Bye. उद्धवः तत्र श्रीविजयो भवति ध्रुवा नीतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिशन्दनसिद्धिं ब्रह्मेशानजनार्दनाः स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं नवजं नित्यं भजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषामङ्गलं येषां हृदिस्थो भगवान् मङ्गलाय तनो हरिः। मङ्गलं भगवान् विष्णुर्मङ्गलं मधुसूदनः मङ्गलं देवकीपुत्रो मङ्गलं गरुडध्वजः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। पूर्णेन्दुप्रतिमद्युतिं निजवदनं शैलं सुताराप्रभां भक्तानां कृपया कराब्जलसद्दिव्यायै संयतां गौरारिग्रहभूतभीमाः सर्वाशुभालक्षणासम्भृत्याशुतिष्ठतामिह महालक्ष्मीं भावये। हरशम्भो महादेव विश्वेशामरवल्लभ शिवशङ्कर सर्वात्मन् नीलकण्ठ नमोऽस्तुते। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। सहस्रशीर्षं जगदेककुण्डलं पीताम्बरं धूम्रसहस्रलोचनम् उदारवीर्यं विशदं श्रगानं नमाम्यनन्तं भुवनैकनाथम्। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेन्द्रियगं स्मरामि। ಪ್ರತಿ ಸತ್ಕರ್ಮ ಮಲ್ಪೊಡ್ದು ಮದ ನಮ್ಮ ಸುರೂಪು ದೇವರ ಪ್ರಾರ್ಥನೆ ಮಲ್ತದು ಅವೆಡ್ದು ಬೊಕ್ಕ ಆ ಬೇರೆ ನಮ್ಮ ಸುರು ನಮ್ಮ ಹಿರಿಯರ ನಮಗೆ ಸಂಪ್ರದಾಯ ದಾಯೇಕ ಪಂಡ ಒಂದು ಅಣ್ಣ ನಮ್ಮ ಸುರುಮಲ್ತಿನಂಚಿತ್ತಿನ ಬೇಲೆ ಅವು ಒವ್ವೇ ಒಂಜಿ ವಿಘ್ನ ಬರಂದೆ ಅವು ಪೊರ್ಲು ಕಡೆಮುಟ್ಟೋಡು ಪಂಡಿನಂಚಿತ್ತಿನ ಒಂಜಿ ಉದ್ದೇಶ. ನನೊಂಜಿ ದಾದ ಪಂಡ ಒಂದು ಅಣ್ಣ ನಮ್ಮ ಬೇಲೆ ಮಲ್ಪರೆ ಪಿತಾಜ್ಞೆ ಪಿರಾದ ಉದ್ದೇಶ ಉಂಡು ಉಂದಲ್ಲ ಪ್ರಯೋಜನಮನುದ್ದಿಶ್ಯ ನಮಂದೋಪಿ ಪ್ರವರ್ತತೆ ಪಂಡಿಲಕ್ಕನೆ ದಾದಾಂಡಲ ಒಂಜಿ ಪ್ರಯೋಜನ ದಾಂತೆ ಏರ್ಲ ಒಂಜಿ ಬೇಲೆ ಮಲ್ಪರೆ ಪಿದಾಡು ಜೆಲ್ಲ ದಾದಾಂಡಲ ಒಂಜಿ ಉದ್ದೇಶ ಉಂಡು. ಅಂಚನೆ ನಮ್ಮಲ ಈ ಮಲ್ಲೋ ಉದ್ದೇಶದಾದ ಪಂಡ ನಮ್ಮ ಇಡೀ ಈ ಜಾಗದ ಭಕ್ತನಗರೆ ಮಾತೆರೆಗೆ ಎಡ್ಡೆ ಆವಡು ಕ್ಷೇತ್ರದ ಸಾನ್ನಿಧ್ಯ ವೃದ್ಧಿ ಆವಡು ಇಡೀ ಭಕ್ತಿನಗರೆ ಮಾತೆರೆಗಲ ಆ ದೇವಿನ ಪೂರ್ಣ ಅನುಗ್ರಹ ಸಿದ್ಧಿ ಆವಡು ಪಂಪಿನಂಚಿತ್ತಿನ ಮಲ್ಲ ಉದ್ದೇಶದಿಯೊಂದು ನಮ್ಮ ಏನಿದೆ ಒಂದು ಚಂಡಿಕಾಯಾಗನು ಆ ದೇವಿ ಅರ್ಪಣೆ ಮಲ್ಪರೆ ನಮ್ಮ ಪಿದಾಡ ಚಂಡಿಕಾಯಾಗ ಪಂಡ ಅಂಡ 700 ಮಂತ್ರ ಉಂಟು. ಆ 700 ಮಂತ್ರವು ಪ್ರತಿಯೊಂದು ಮಂತ್ರಲ ದೇವಿನ ಮಹಿಮೆ ಪಂಡ ಒಂಜಿ ಕಾಲವು ಮಹಿಷಾಸುರೆ ಅಂಚನೆ ಶುಂಭನಿಶುಂಭೆರು ಮಧುಕೈಟಬೇರು ಮಾತ ಸಂಹಾರ ಮಂತುದು ದೇವಾದಿ ದೇವಗಣಗಳೇ ಕೂಡ ಅಗಲೆಗೆ ಓಡಿತ್ತನಂಚಿತ್ತಿನ ಸ್ಥಾನನು ಕೊಡ್ತಿನಂಚಿತ್ತಿನ ಆ ಮಹಾತಾಯಿ ಅಂಚಿತ್ತಿನ ಆ ದೇವಿನ ನಮ್ಮ ಎನಿಸಿದ ನೋಟ ನಮ್ಮ ಆರಾಧನೆ ಮಲ್ಪರೆಗುಲ್ಲ ಆ ದೇವಿ ಆ ಕೊಡ್ತಿನಂಚಿತ್ತಿನ ಆಹುತಿನ ಸಹಸ್ರೋಪಾದರೆ ಸ್ವೀಕಾರ ಮಾಡ್ಕೊಂಡು ನಮ್ಮ ಇಡೀ ನಮ್ಮ ಭಕ್ತಿಯರ್ನಗಡೆ ಮಾತರೆಗಳ ಬರ್ತಿನಂಚಿತ್ತಿನ ದಾದಾಂಡದ ಒಂಜಿ ತೊಂದರೆನ ಆಪತ್ತುಲ ಕಷ್ಟ ನಷ್ಟ ಇತ್ತನೊಂದಾಂಡ ಅವೇನು ಪೂರ ಪರಿಹಾರ ನಾವು ಕೊರದು ಮುಖ್ಯವಾದ ದುರ್ಗೆನ ಅನುಗ್ರಹ ಇತ್ತನೊಂದಾಂಡ ನಮಕ್ ಜೀವನೋಡು ಓಡಿತ್ತನಂಚಿತ್ತನ ಮಲ್ಲು ಸುಖದಾದ ಆರೋಗ್ಯಲ ಆಯುಷ್ಯಲ ಅವೇನೇ ಆ ದೇವಿ ಚಂಡೀ ಕವಚಡು ಪನ್ನಗ ಜೀವೇದ್ ವರ್ಷಶತಂ ಸಾಗ್ರಂ ಅಪಮೃತ್ಯು ವಿವರ್ಜಿತ ನಶ್ಯಂತಿ ವ್ಯಾಧಯ ಸರ್ವೇ ಲೂತಾ ವಿಸ್ಫೋಟಕಾದಯ ಪನ್ನೊಂದಾಂಡ ಈ ದೇವಿನ ಆರಾಧನೆ ಮಲ್ತನೊಂದಾಂಡ ಚಂಡಿಕಾ ಯಾಗ ಮಲ್ತಾಂದಾಂಡ ಮಾತ ಭಕ್ತರೆಗಳ ಬರ್ಪಿನಂಚಿತ್ತನ ತೊಂದರೆ ಪೂರ ನಿವೃತ್ತಿಯಾಗ ಆತ ಮಾತ್ರ ಬಂದೆ ಜೀವೇದ್ ವರ್ಷ ಶತಂ ಈ 100 ವರ್ಷ ಮುನ್ನೂರು ಜೀವನ ಮಲ್ಪರೆ ಓಡಿತನಂಚಿತ್ತನ ಸುಖನು ಆ ಮಹಾದಾಯ ಅನುಗ್ರಹ ಮಲ್ತು ನನಗೆ ಇಂಕ ಬಣ್ಣಂದಾಂಡ ಅಪಮೃತ್ಯು ವಿವರ್ಜಿತ ಒವ್ವೇ ಒಂಜಿ ಅಪಮೃತ್ಯು ದಾಲ ಬರಂದೆ ಪೊರ್ಲುಡು 100 ವರ್ಷ ಅನುಭವಿಪರೆಗೆ ಓಡಿತನಂಚಿತ್ತನ ಆಯುಷ್ಯನು ಆ ಮಹಾದಾಯ ಅನುಗ್ರಹ ಮಲ್ಪು ಆತ ಮಾತ್ರ ಬಂದೆ ನಶ್ಯಂತಿ ವ್ಯಾಧಯಸ್ಸರ್ವೇ ಲೂತಾ ವಿಸ್ಫೋಟಕಾದಯ ನನ್ನ ಬರ್ಪಿನಂಚಿತ್ತನ ದಾದಾಂಡ ಒಂಜಿ ರೋಗಲು ಇತ್ತನಂದಾಂಡ ರೋಗವು ಕಾರಣ ಆಯನಂಚಿತ್ತನ ದುರಿತನು ಪೂರ ಪರಿಹಾರ ಮಲ್ತು ರೋಗನು ಪರಿಹಾರ ಮಲ್ಪನ ಮುಖಾಂತರವಾದ ನಮಗೆ ಬೋಡಿತ್ತಿನಂಚಿತ್ತನ ಆರೋಗ್ಯನು ಆ ಮಹಾತಾಯಿ ಅನುಗ್ರಹ ಮಲ್ಪುದು ಜೀವನದ ಆರೋಗ್ಯದ ಆಯುಷ್ಯನ ಒಂದು ರಡ್ಡು ಸಂಪತ್ತು ನಮ್ಮಟ ಇತ್ತನಂದಾಂಡ ఒక ಮನುಷ್ಯ ಪ್ರಯತ್ನದಾವ ನಮ್ಮ ಏತ್ಲ ಈ ಎತ್ತರದ ಸ್ಥಾನವನ್ನು ನಮ್ಮ ಹೊಂದೋಲಿಲ್ಲ ಏಕ ಬೋಡಿತ್ತನಂಚಿತ್ತನ ಸಾಧನೆ ನಾವು ಮಲ್ಪೊಲಿಲ್ಲ ಅನ್ನೆಡ್ದವರ ಆ ರಡ್ಡು ಸಂಪತ್ತನ್ನು ಮುಖ್ಯವಾದ ಆ ಮಹಾತಾಯಿ ಅನುಗ್ರಹ ಮಲ್ಪು ಅಂಚಿತ್ತಿನ ಆ ಚಂಡಿಕಾಯಾಗನು ನಮ್ಮ ಇಲ್ಲದ ನೋಡು ದೇವಿಗೆ ಅರ್ಪಣೆ ಮಲ್ತೊಂದುಲ್ಲ ದೇವಿಯನ್ನು ಸಂತೋಷದ ಸ್ವೀಕಾರ ಮಲ್ತೊಂದು ಕ್ಷೇತ್ರದ ಸಾನ್ನಿಧ್ಯ ವೃದ್ಧಿಯಾವು ಈ ಜಾಗದ. ಮಾತ ಭಕ್ತರನ್ನಗಲ ಬತ್ತದು ದೇವಿನ ಆರಾಧನೆ ಮಲ್ಪುನಂಚಿತ್ತಿನ ಯೋಗ ಭಾಗ್ಯ ಮಾತೆರೆಗ್ಲ ಅನುಗ್ರಹ ಮಲ್ಪು ಇಡೀ ನಮ್ಮ ಒಂಜಿ ಪರಿವಾರವು ಇಡೀ ಒಂಜಿ ನಮ್ಮ ಭಕ್ತವರ್ಗವು ಮಾತೆರೆಗ್ಲ ಬೋಡಿತ್ತಿನಂಚಿತ್ತಿನ ಶ್ರೇಯಸ್ಸನ್ನು ಅಂಚನೆ ಆರೋಗ್ಯ ದೀರ್ಘಾಯುಷ್ಯ ಮನಸ್ಸಿಗೆ ಬೋಡಿತ್ತಿನಂಚಿತ್ತಿನ ನೆಮ್ಮದಿ ಅಂಚನೆ ಅಗಲಗಲ ವೃತ್ತಿಡು ಬೋಡಿತ್ತಿನಂಚಿತ್ತಿನ ಯಶಸ್ಸನ್ನು ಸಮಾಜದ ಎಡ್ಡೆ ಸ್ಥಾನಮಾನ ಗೌರವನ ಪೂರ ಆ ಮಹಾತಾಯಿ ಪರಮಾನುಗ್ರಹ ಮಲ್ತದ್ದು ನಡಪುಡಡು ಪಂಡದು ದೇವಿಡ ಪ್ರಾರ್ಥನೆ. विपरीतमतिप्रभूतवादानिरस्य कृतवान् भुवि तत्त्ववादं सर्वेश्वरो हरिरति प्रतिपादयन्। पर्यन्तम् आनन्दतीर्थमुनिवर्यमहं नमामि। वृत्तित्वयार्ता लोकादेवी त्वं विष्णुना धृता त्वञ्च धारय मां देववितरं गुरुजासनम्। अपसर्पन्तु ते भूता ये भूता विसंस्थिता ये भूता विघ्नकर्तारः तेन शन्तु शिवाज्ञया। भूतप्रेतपिशाचा ये चान्ये भुवि बारका तेषामपेरोधेन ब्रह्मकर्मसमारभे निरस्तपरावसुः इदमहमर्वासोः सदने सीदामि। स्वस्ति गङ्गाद्या सर्वतीर्थाभिमानि देवतात्र सन्निहिता सन्तो। कृष्ण कृष्ण गोविन्द गोविन्द विष्णोराज्ञया प्रवर्तमानस्य आद्यब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणपार्श्वे दण्डकारण्ये गोदावर्याः दक्षिणकूले शालिवानशके बुद्धावतारे परशुरामक्षेत्रे अस्मिन् वर्षे वर्तमाने विवारिके विश्वावसुनाम संवत्सरस्य दक्षिणायणे शरदृतौ कन्यारिके आश्वयुजमासे शुक्लपक्षे नवम्यां पुण्यतिथौ वासरः सौम्यवासरयुक्तायां शुभतिथि शुभवार शुभनक्षत्र शुभयोग शुभकरणादेवं गुणविशेषणविशिष्टायां शुभपुण्यतिथौ अस्मदादिगुरूणां श्रीमन्मध्वाचार्याणां हृत्कमलमध्यनिवासि वासुदेवसङ्कर्षण प्रद्युम्नानिरुद्ध चतुर्मूर्त्यादिनन्तावतारात्मकश्री महाकाली महालक्ष्मी महासरस्वत्यात्मक चण्डिका दुर्गान्तर्गत लक्ष्मीनरसिंहप्रेरणया लक्ष्मीनरसिंहप्रीत्यर्थम् अस्य यजमानस्य नक्षत्रे वृषभराशौ जातायाः कवननाम्न्याः ये ग्रहारिष्टस्थानेषु स्थिताः तेषां ग्रहाणां सकाशात् शुभैकादशस्थानप्राप्त्यर्थं तयोः दम्पत्योः यजमानस्य सर्वेषां सह कुटुम्बानां क्षेमस्थैर्वीरविजयाभ्याैरारोग्यानन्दैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्यचतुर्विधपुण्यपुरुषार्थसिद्ध्यर्थम् आध्यात्मिकादिदैविका आदिभौतिकाख्यनवनवजनिततापत्रयनिवृत्त्यर्थं राजभया चोरभया अग्निभया विषभया सर्पभया शत्रुभया शृङ्गिभया पतनभयादिसमस्तभयनिवारणार्थं मृत्यु अपमृत्यु व्याळमृत्यु घोरमृत्यु दुष्टमृत्यु क्षुद्रमृत्यु कालमृत्यु कण्टकमृत्यु पैशाचमृत्युयादि सप्तविधमृत्युपीडापरिहारार्थं परीकृता स्तम्भनमोहनविद्वेषण आकर्षण परमन्त्रयन्त्र कृत्रिमविषचूर्ण भस्मचूर्णाभिचारकृत्रिमाय समस्तबाधानिरसनार्थं सर्वापच्छान्तिपूर्वक विपुलधनधान्य सन्ततिवृद्धि स्थिरलक्ष्मी कीर्तिलाभ शत्रुपराजयादि सदाभीष्टार्थसिद्ध्यर्थम् आरोग्यपूर्णदीर्घायुष्याभिवृद्ध्यर्थं विशेषतः व्यवहारक्षेत्रे सर्वथा अभिवृद्ध्यर्थं सर्वतः जयसिद्ध्यर्थम् अलक्ष्मीनिवारणपूर्वक लक्ष्म्यातिरत्वप्राप्त्यर्थं विशेषतः चण्डिका महाकाली दुर्गाकोपशापनिवारणपूर्वक दुर्गानुग्रहप्रसादसिद्ध्यर्थं विशेषतः महाकाली महालक्ष्मी महासरस्वत्यात्मका चण्डिका दुर्गान्तर्गतलक्ष्मीनृसिंहस्य रक्षाप्रसादसिद्धिद्वारा समस्तभक्तजनानां चिन्तितमनोभीष्टार्थसिद्ध्यर्थम् अद्य आचार्यमुखेन सर्वप्रायश्चित्तरूप चण्डिका होमाख्यम् आचार्यमुखेन कर्म कारयिष्ये। निर्विघ्नेन परिसमाप्त्यर्थम् आदौ श्रीगुरुगणेशप्रार्थनं करिष्ये। प्रत्ययमण्डलमध्यस्थाः पूर्णबोधमतानुगा विष्णुहृदया तान् नमस्ते गुरुन् मम श्रीगुरुभ्यो नमः। प्रार्थनां समर्पयामि। गुरुकुले मनस्सु स्मरणे मल्तुण्णे श्रीगुरुभ्यो नमः। प्रार्थनां समर्पयामि। अनुज्ञां देहि। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य निजायते। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नच्छिदे तस्मै गणाधिपतये नमः। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। महागणपतये नमः। क्षिप्रप्रसादाय नमः। प्रार्थनां समर्पयामि। महागणपति देवरಡ ಪ್ರಾರ್ಥನೆ ಮಲ್ಪಲೆ। ಮಲ್ಪಿನ ಸತ್ಕರ್ಮನಿ ನಿರ್ವಿಘ್ನವಾದಿ ನೆರವೇರಿಸಾಕೊರದು ಮಾತ ರೀತಿಯ ತೊಂದರೆಗಳು ದುರ್ಗಾ ಕೋಪ ಶಾಪಗಳು ಅಥವಾ ಇವೇ ರೀತಿಯ ಸಮಸ್ಯೆಗಳಿತ್ತು ಮಾತ ಮಹಾಗಣಪತಿ ದೇವರ ಮಾತು ವಿಶೇಷವಾದ ಪರಿಹಾರ ಮಾತ ಮಲ್ಪಾಗೊರದು ಮಲ್ಪಿನ ಸತ್ಕರ್ಮದ ಸತ್ಪುಣ್ಯ ಫಲ ಇಂಕ್ಲೆ ಕುಟುಂಬಸ್ಥೆರಗಳ ಅಂಚನೆ ಈ ಗ್ರಾಮಗೂ ಸೇರಿದ ಮಾತ ಜನಕುಲೆಗ ದೇವರ ಅನುಗ್ರಹ ಮಲ್ತದು ಉತ್ತರೋತ್ತರ ಶ್ರೇಯಸ್ಸು ಮಲ್ಪಾಕೊರಡು ಬಂದು ಮಹಾಗಣಪತಿ ದೇವರ ಭಕ್ತಿಡ್ಲ ಶ್ರದ್ಧೆಡ್ಲ ಪ್ರಾರ್ಥನೆ ಮಲ್ತುಂಡು. ಮಹಾಗಣಪತೇ ನಮಃ. ಕ್ಷಿಪ್ರಪ್ರಸಾದಾಯ ನಮಃ. ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ. ಕರ್ಮಾವಸಾನಪರ್ಯಂತಂ ನಿರ್ವಿಘ್ನಂ ಕುರು ನಿರ್ವಿಘ್ನಂ ಕುರು ನಿರ್ವಿಘ್ನಂ ಕುರು. ಆಚಾರ್ಯಸ್ತು ಯಥಾ ಸ್ವರ್ಗೇ ಶಕ್ರಾದೀನಾಂ ಬೃಹಸ್ಪತಿಃ ತಥಾ ತ್ವಂ ಮಮ ಪೂಜೆಯಸ್ಮಿನ್ ಆಚಾರ್ಯೋ ಭವ ಸುವ್ರತ. ಅವಡ ನಿಗಳ ಉದ್ದೇಶವಾದ ಮಾತ ಆ ಭಟ್ರನಕಲದ ಮಾತ ಬರ್ರೆ ಬಂಡದ ಅಕಲದ ಮಾತ ಆ ಸತ್ಕರ್ಮನಿ ಮಾತ ಮಲ್ಪಾಂದುಲ್ಲರ್ ಅಪನ ಮಲ್ಪಿನ ಸತ್ಕರ್ಮ ಪೂರ ದೇವರನ್ನ ಚಿತ್ತಕ್ಕೂ ಬರಡು ಮಾತ ರೀತಿದ ಇವೇ ರೀತಿದ ಸಮಸ್ಯೆಗಳು ಬಾಧೆಗಳು ದೋಷಗಳು ಅಥವಾ ಇವೇ ರೀತಿದ ಆ ದುರ್ಗಾ ಕೋಪ ಶಾಪಳು ಮಾತ ಇತ್ತನಲ್ಲವನಿ ಮಾತ ಆ ಮಹಾತಾಯಿ ಮಾತ ಪರಿಹಾರ ಮಾತ ಮಲ್ಪಾಕೊರ್ದು ಇನಿ ನಡಪಾಕೊರ್ಪಣಿ ಆ ಚಂಡಿಕಾ ಯಾಗದ ಸತ್ಪುಣ್ಯ ಫಲ ಕುಟುಂಬಸ್ಥೆರಗಲ ಅಂಚನೆ ಈ ಗ್ರಾಮ ರಾಷ್ಟ್ರಗಳ ದೇವರ ಅನುಗ್ರಹ ಮಲ್ತದು ಮಾತೆರನೆಲ್ಲ ಉದ್ಧಾರ ಮಲ್ತು ನಡಪಾಕೊರಡು ಪಂದು ವಿಶೇಷವಾದ ದೇವರ ಪ್ರಾರ್ಥನೆ ಮಲ್ತೊನ್ನೆ ಅಂಚನೆ ಎಂಕುಳಿನ ಗುರುಪದೇಶ ಇತಿ ಪ್ರಕಾರವಾದ ಆ ಸತ್ಕರ್ಮನಿ ಮಾತ ಮಲ್ಪಾಕೊರದು ಐತ ಪುಣ್ಯಾಂಶ ದಾನಿ ಮಾತ ಉಂಡೋ ಪೂರ ನಿಗಳಿಗೆ ದೇವರ ಅನುಗ್ರಹ ಮಲ್ತದು ಈ ಕ್ಷೇತ್ರ ಬೆಳಗುಲಕ ಮಹಾತಾಯಿನ ಪರಿಪೂರ್ಣ ಅನುಗ್ರಹ ರಕ್ಷಣೆಗಳ ಪ್ರಾಪ್ತಿ ಆವಡ ಪಂದು ಎಂಕುಳು ದೇವರ ಪ್ರಾರ್ಥನೆ ಮಲ್ತೊಂದು ಕರ್ಮನಿ ಆರಂಭ ಮಲ್ತೊಂದುಲ್ಲ. ಯಥಾ ಜ್ಞಾನತಃ ಕರ್ಮ ಕರಿಷ್ಯಾಮಃ ತತ್ತಸ್ಥಾನೇ ತಿಕ್ತ್ವಾ ಕರ್ಮ ಸಾಂಗತಾಂ ಕುರ್ಯುಃ. हरिः ॐ। ॐ स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यदीतिरनर्वणाः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुमुपब्रवामहे सोमं स्वस्ति भुवानस्य यस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः। विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निस्वस्तये देवा आवन्द्रभवस्वस्तये स्वस्ति नो रुद्रपात्वं हासः स्वस्ति मित्रावरुणा स्वस्ति पथ्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति पन्था मनोचरेम सूर्या चन्द्रमसा आविव पुनर्ददता ज्ञाता जानता सङ्गामेमहि स्वस्तयानं तार्क्ष्यमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरग्नमिन्द्रा सकं समत्सो बृहद्यशो नावामिहारूहेम अंहो मुचा माङ्गिरा सङ्गयं च स्वस्त्यात्रेयं मनसा च तार्क्ष्यम् प्रयातवाणिच्चरणं प्रपद्ये स्वस्ति संबाधे स्वभायन्नो अस्तु। ॐ प्रातरग्निं प्रातरिन्द्रं भवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्माणस्पतिं प्रातः सोममुतरुद्रं भुवेम। प्रातर्जितं भगामुग्रं भूवेम वयं पुत्रमदितेर्यो विधर्ता आर्द्रश्चिद्यं मन्यामानस्तुरश्चिद्राजा चिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्याराधो भगे मां दियमुदावाददन्नः भगप्रणो जनय गोभिरश्वै भगप्रनिर्भृन्नृवन्तस्याम उतेदानीं भगावन्तस्यामोत प्रपित्त उत मध्ये अह्नाम् उतोदिता मघवन्सूर्यस्य वयं देवानां सुमतो स्याम भगा एव भगावाङ्गत्तु देवास्तेन वयं भगावन्तस्याम तन्त्वा भग सर्व इज्जो हवेति सनो भगपुर एता भावेह समध्वरा योषसो नमन्ददधिक्रावे एव शुचाये पदाय अर्वाचीनं वातुविदं भगन्नो रतामिवाच्वा वाजिन आवाहन्तो अश्वावतीर्गोमातेर्नौषासो वीरवातीः सदा मुच्छन्तु भद्राः घृतं दुहाना विच्युतप्रपीता यूयं पातस्त्वत्तिभिः सदा नः। ॐ ॐ सं समिद्युवसे वृषन्नग्ने विश्वान्यर्य इळस्पदे समिध्यसे स नो वसोऽन्यापारां सङ्गच्छध्वं संवादध्वं सम्भो मनां त्रिजानतां देवा भागय्यता पूर्वे सञ्जानाना उपासाते समानो मन्त्रः समेतिस्तमानी समानं मनः सह चित्तमेषाम् समानं मन्त्रामभिमन्त्र एव समानेनावो हविषा जुहोमि समानीव आकोतिः समानार्दायानिवः समानवस्तु वो मनो यथा आवत्तु सह साति। ॐ ॐ अर्गलं कीलकं चादो पठित्वा कवचं पठे जपे सप्तशतीं पश्चात् क्रमये शशिवोदितः अर्गलं दुरितं हन्ति कीलकं पददं तथा कवचं रक्ष्यते नित्यं चण्डिका तृतयं जपेत् अर्गलं हृदये स्थितता नर्गलवानसो भविष्यतीति निश्चित्य शिवेन रचितं पुरा कीलकं हृदये स्थितस्य सर्वे मनोरथाः भविष्यन्ति न सन्देहो नान्यथा शिवभाषितं कवचं हृदयस्य सवज्रकवचकलो ब्रह्मणा निर्मितं पूर्वम् इति निश्चित्य एव वा अर्गलं पापनाशं च दारिद्र्यस्य तथार्गलम् इदमादौ पठित्वा तु पश्चात् श्रीचण्डिकां जपेत्। अस्य श्री अर्गलास्तोत्रमहामन्त्रस्य स्वर्णाकर्ष्णभैरवर्षिः अनुष्टुप्छन्दः श्रीमहाकाली देवता आं बीजं गं शक्तिः लं कीलकं श्रीचण्डिका प्रसादसिद्ध्यर्थे पारायणे विनियोगः। ॐ आं हृदयाय नमः। ॐ गं जरदे स्वाहा। ॐ लं शिखायै वषट्। ॐ आं कवचाय हुं। ॐ गं नेतत्रयाय वौषट्। ॐ लं अस्त्राय पट। ॐ भूर्भुवस्वरोम् इति दिग्बन्धः। ध्यानं प्रकाशमध्यस्ति चतिस्वरूपां वराभये सन्दतीं त्रिनेत्रां सिन्दूरवर्णामतिकोमङ्गलाङ्गीं मायामयीं तत्त्वमयीं नमामि। ॐ ह्रीं श्रीं आं गं लं सर्वजनसम्मोहिन्यै चण्डिकायै नमः। ॐ नमश्चण्डिकायै। जय त्वं देवि चामुण्डे जय भूतापहारिणि जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। ॐ नमश्चण्डिकायै। ॐ जयन्ते मङ्गलाकाले भद्रकाले कपालिनी दुर्गा क्षमा शिवा धात्री सुधा स्वाहा नमोऽस्तु ते। मधुकैटपविद्राविविधातृवरदे नमः। रूपं देहि जयं देशो देहि द्विषो जहि महिषासुरसेनान्ते महिषासुरमर्दिनी रूपं देहि जयं देशो देहि द्विषो जहि वन्दिताङ्घ्रगे देवि सर्वसौभाग्यदायिनी रूपं देहि जयं देशो देहि द्विषो जहि चण्डिके सततं विद्धे जयं दास्यसि भक्तितः रूपं देहि जयं देशो देहि द्विषो जहि अनन्तरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देशो देहि द्विषो जहि सुधूम्रलोचनमदे चण्डमुण्डविनाशिनी रूपं देहि जयं देशो देहि द्विषो जहि रक्तबीजवदे देवी महाकाली नमोऽस्तुते। रूपं देहि जयं देशो देहि द्विषो जहि निशुम्भहन्त्रे देवेशु शुम्भासुरविमर्दिनी। रूपं देहि जयं देशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वां तां चण्डिके व्याधिनाशिनीं। रूपं देहि जयं देशो देहि द्विषो जहि चण्डिके सततं ये त्वामर्चयन्ति इह भक्तितः। रूपं देहि जयं देशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि देवि परं सुखं। रूपं देहि जयं देशो देहि द्विषो जहि विदेहि द्विषतां नाशं विदेहि बलमुच्चकैः। रूपं देहि जयं देशो देहि द्विषो जहि विदेहि देवि कल्याणं विदेहि पुलां श्रियं। रूपं देहि जयं देशो देहि द्विषो जहि विद्यावन्तं विषत्वन्तं लक्ष्मीवन्तं च मां कुरु। रूपं देहि जयं देशो देहि द्विषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपं देहि जयं देशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्रसंस्तुते परमेश्वरी। रूपं देहि जयं देशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या त्वम्बिके। रूपं देहि जयं देशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी। रूपं देहि जयं देशो देहि द्विषो जहि सुरासुरशिरोरत्ननिर्गृष्टचरणेमिके। रूपं देहि जयं देशो देहि द्विषो जहि इन्द्राणीपतिसद्भावपूजिते परमेश्वरी। रूपं देहि जयं देशो देहि द्विषो जहि देवि प्रचण्डदोर्दण्डदैत्यदर्पविनाशिनी। रूपं देहि जयं देशो देहि द्विषो जहि देवि भक्तजनोद्दामदत्तानन्दोदयम्बिके। रूपं देहि जयं देशो देहि द्विषो जहि पुत्रां देहि धनं देहि सर्वकामां च देहि मे। रूपं देहि जयं देशो देहि द्विषो जहि पत्नी मनोरमां देहि मनोवृत्तानुतारिणीं तारिणीं दुःखसंसारसागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती सङ्ख्या फलमाप्नोति नित्यशः। इति मार्कण्डेयपुराणे अर्गलास्तोत्रं सम्पूर्णम्। अस्य श्रीदेवीकीलकस्तोत्रमहामन्त्रस्य विशुद्धज्ञानऋषि अनुष्टुप्छन्दा श्रीमहालक्ष्मीर्देवता क्लां बीजं क्लीं शक्ति क्लूं कीलकं श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे पारायणे विनियोगः। ॐ क्लां हृदयाय नमः। ॐ क्लीं हृदये स्वाहा। ॐ क्लौं शिखायै वषट्। ॐ क्लीं कवचाय हुं। ॐ क्लौं नीतत्रयाय वषट्। ॐ क्लहस्त्रापिटों भूर्भुवस्सुरोमिति दिग्बन्धः ध्यानम्। शोणप्रभं सोमकलावतं तं पाणिस्फुरत्पञ्चचरेक्षुचापं प्राणप्रियं नौमि पिनाकपाणे कोणस्त्रयस्तं कुलदैवतं मे। ॐ ह्रीं श्रीं क्लीं आं गं लं सर्वजनसम्मोहिनी चण्डिकायै नमः। ॐ नमश्चण्डिकायै। ॐ जयत्वं देवि चामुण्डे जयभूतापहारिणी जय सर्वगते देवि कालरात्रि नमोऽस्तु ते। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वमेतद्विनायन्तु मन्त्राणामपि कीलकं सोऽपि क्षेमं वाप्नोति सततं जाप्यतत्परः। सिद्ध्यन्त्युच्चाटनादीनि कार्याणि सकलान्यपि अनेन स्तुवतों देवीं स्तोत्रमन्त्रेण नित्यशः। न मन्त्रो नोचितं तस्य न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः। कृत्वा निमन्त्रयामास सर्वमेदं विदं शुभं स्तोत्रं वै चण्डिकायास्तु यच्च गुह्यं चकारसः। समाप्तिर्नस्य पुण्यस्य तामितामन्नियन्त्रणां सोऽपि क्षेमं वाप्नोति सर्वमेव न संशयः। कृष्णाष्टम्यां चतुर्दश्यां नवम्यां वा समाहितः ददाति प्रतिगृह्णाति नानतेषा प्रसीदति। इत्थं रूपेण केलेन महादेवेन कीलितं यो निष्कैलामिदायीनं नित्यं जपति सुस्फुटं। ससिद्धः सकणस्सोऽपि गन्धर्वो जायते वने नैवापदमवाप्नोति भयं क्वापि हि जायते। नापमृत्युभयं तस्य मृतो मोक्षं अवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत हि कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्बन्धम् इदं प्रारभ्यते बुधैः। सौभाग्याति चेत् दृश्यते तत्सर्वं तत्प्रसादेन तेन जाप्यविदं शुभं। शनैः जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यते भवत्येव समग्रापि ततः प्रारभ्य मे वदत। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिपरो मोक्षस्तूयते सा न किञ्जनैः। इति कीलकस्तोत्रं सम्पूर्णम्। अस्य श्रीसप्तशतिका देवी कवचस्तोत्रमहामन्त्रस्य मार्कण्डेय ऋषि अनुष्टुप्छन्दा शक्तित्रयस्वरूपिणी महारूपिणी भगवती दुर्गाख्या श्रीमहाकाली महालक्ष्मी महासरस्वती देवता रां बीजं ह्रीं शक्तिः रों कीलकम् इष्टकाम्यार्थसिद्ध्यर्थे पारायणे विनियोगः। ओम शं तेजोज्वालामानिपावके ओम रामनन्दाय हृदयाय नमः। ओम शं तेजोज्वालामानिपावके ह्रीं रक्तदन्तिकाय हृदये स्वाहा। ओम शं तेजोज्वालामानिपावके ओम रूं शाकम्भरी शिखायै वषट्। ओम शं तेजोज्वालामानिपावके ओम ह्रीं भीमाय कवचाय हुं। ओम शं तेजोज्वालामानिपावके ओम रौं भ्रामरी नितत्रयाय वषट्। ओम शं तेजोज्वालामानिपावके ओम रः शवदूते अस्त्राय पट। ओम भूर्भुवस्सुरोमिति दिग्बन्धः ध्यानम्। शङ्खं चर्मधनुशरं च दधतीं बिभ्रामितां तर्जनीं सव्ये चक्रमसिं महेशमितरे त्रय्यत्रिशूलं भुजैः सन्नद्धां विविधायुधैः परिवृतां मन्त्रे कुमारी धनैः ध्यायेदिष्टवरप्रदां त्रिनयनां सिंहादिरूढां शिवाम्। ॐ ह्रीं श्रीं क्लीं आं गं लं सर्वजनसम्मोहिनी चण्डिकायै नमः। ॐ नमः चण्डिकायै। ॐ जयत्वं देवि चामुण्डे जय भूतापहारिणि जय सर्वगते देवि कालरात्रि नमोऽस्तुते। ॐ नमः चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरनृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं वस्तु सर्वलोकोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्रेति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रकण्ठेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रि च महागौरीति चाष्टमं नवमं देवदूती च नवदुर्गा प्रकीर्तिताः। उक्तानेतानि नामानि ब्रह्मणैव महात्मना। इदं भक्तिमते देयं न भक्ताय कदाचन नास्तिकाय च दुष्टाय कृतघ्नाय चतायिने अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ता शरणं गताः। न तेषां जायते किञ्चित् अशुभं रणसङ्कटे आपदं तेषु पश्यामि शोकदुःखभयं नहि। येस्तु भक्त्या तु तानूनं तेषां सिद्धिः प्रजायते। प्रेतसंता तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोपशोभिताः नानावस्त्रपरिधाना नानागन्धानुलेपनाः मौक्तिकेतुशुभैर्दिव्यहारनूपुरकुण्डलैः इन्द्रनीलै महानीलै पद्मरागैश्च शोभिताः दृश्यन्ते रथमारूढा देव्यक्रोधसमन्विताः। शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं केटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं च वज्रं च शार्ङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानि तं देवानां च हिताय वै। महाबले महामाये महाभयविनाशिने त्राहि मां देवि दुष्प्रेक्ष्य शत्रूणां भयवर्धिनि। लक्ष्मीं पद्मासना पद्मा पद्महस्तामरिप्रियां श्वेतरूपधरां देवीं मित्वाभरणभूषितां मूलदेवी परिवृता स्थिता सर्वत्र मातरः। सर्वदुःखप्रशमनीं देवीं हृदयसंस्थितां नानावश्येषु विच्छिन्नां नानामङ्गलशोभितां सूर्यकान्तिसमायुक्तां चन्द्रकान्तिसमप्रभां दिव्यसिंहासने देवी विमाने च शोभिते आरोग्यभूषितां देवीं कुण्डलाङ्गदकङ्कणैः। सारथिस्तु भवेद्ब्रह्मा चान्महेशस्तथायुधं विष्णुरात्मानुगा सर्वे रत्यादद्या मनोरथं प्राच्यां रक्षतु मामेन्द्रियाग्नेयामग्निदेवता दक्षिणे वतु वाराही नैऋत्यां खड्गधारिणीं प्रतीच्यां वारुणी रक्ष्यतु वायव्यां मृगवाहिनीं उदीच्यां पातु कुबेरी ईशान्यां शूलधारिणीं ऊर्ध्वं ब्रह्माणि मे रक्ष्यतस्तात् वैष्णवी तथा। एवं दशशौ रक्षे चामुण्डा शिववाहनां जया मे अग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे च अपराजिता शिखामुद्योतिनी रक्ष्येतु मामूर्ति व्यवस्थिता मालाधरलाटे च भ्रुवो रक्ष्येत यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये हिमकण्ठा च नासिके शङ्किनी चक्षुषे रक्ष्ये श्रोत्रयोर्विन्ध्यवासिनी कपोलौ कालिका रक्ष्येत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकलजिह्वायां च सरस्वती दन्तां रक्ष्यत गोपेरी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च नमघण्टा च तालुके कामाक्षी च मुखं रक्ष्यत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवं चेदनुर्धरी नीलग्रीवा बहिः कण्ठे नलिका नलकोपरि खड्गधारण्यभो स्कन्दो बाहो मे वज्रधारिणी हस्तयो दण्डिनी रक्ष्येदम्बिका चाङ्गुली सदा नकां चोलेश्वरी रक्ष्येत् कुक्षिं रक्ष्येत् कुलेश्वरी तनो रक्ष्ये महालक्ष्मी मनःशोकविनाशिनी तदे ललिता देवी उदरे शूलधारिणी नाभिं च कामिनी रक्ष्येत् गुह्यं गुह्येश्वरी तथा दुर्गा च मे कुदं रक्ष्यत् कट्यां भगवती तथा भूतानां नायिका मे ड्रोरुमे शिवायिनी जङ्गे महाबला प्रोक्ता जानुमध्ये पिनाकलीं उल्पयोर्नारसिंही च पादौ चामिततेजसे पादाङ्गुलेषु श्रीरक्ष्ये पादादस्थलवासिनी करालिनी पादनकानरोमाण्यपेर्दकेशिनी रोमकोपेषु गोपेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसा न्यस्तिमेधांसि पार्वती। अन्त्राणि कालरात्रि च पित्तञ्च मुकुटेश्वरी पद्मावती पद्मकोशे कपे चूडामणिस्तथा ज्वालामुखी नखज्वाला भेद्या सर्वसन्निशो चक्रं ब्रह्माणि मे रक्षे छायां चत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षे संसारतारिणी प्राणापानौ तथा व्यानं समानो दानमेव च वज्रदंष्ट्रातु मे रक्ष्यति प्राणान् कल्याणशोभना रसं रूपं च गन्धं च शब्दं स्पर्शं च योगिनी सत्त्वं रजस्तमश्चैव रक्षे नारायणी तथा आयुरक्ष्यतु वाराही वर्म रक्ष्यतु शाङ्करी यशकीर्तिं च लक्ष्मीं च सदा रक्ष्यतु वैश्वत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति लीलया परमेश्वर्यमतुलं प्राप्यते भूतले मां निर्भयो जायते मर्त्यसङ्ग्रामेषु पराजितः त्रैलोक्ये तु भवेत् पूजा कवचेनामृतो यः इदं तु देव्या कवचं देवानामपि दुर्लभं यः पठे प्रयतो नित्यं सन्ध्यं श्रद्धयान्वितः देवी कला भवेत् तस्य त्रैलोक्येषु पराजितः जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं वापि कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा केचराश्चैव कुटिलाश्चोपदेशिकाः सहजाकुलजामाला शाकिनी डाकिनी तथा अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला कूष्माण्डा वीरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदिदं च ते मानो नतिर्भवेद् राज्ञस्तेजोवृद्धिः प्रजायते यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले तस्मात् जपे सदा भक्त्या कवचं कामदं मे निर्विघ्नेन भवेत् सिद्धिचण्डी च समुद्भवा यावद्भूमण्डलं दत्ते सशैलवनकानं तावत्तिष्ठति वेदिन्यां सन्तति पुत्रपौत्रके देहान्ते परमं स्थानं यस्तुरैरपि दुर्लभं तत्पदं समाप्नोति यावदा भूतसम्प्लवम्। इदं तु कवचं देव्या लिखितं पुस्तकं गृहे यस्य तिष्ठति वै पूज्यस्य सर्वभयवर्जितः इति वाराहपुराणे हरिहरब्रह्मविरचितं देव्या कवचं सम्पूर्णम्। प्रार्थनं करिष्ये रमापतिं पूर्णगुणं मुकुन्दं व्यासं च विज्ञानसहस्रभानुं पूर्णप्रबोधं च सुतत्त्वदीपं क्रमाद् गुरुंश्च प्रणमामि मूर्ध्ना। श्रीगुरुभ्यो नमः। प्रार्थनां समर्पयामि। रक्तामरो रक्ततनो रक्तमाल्यानुलेपनः महोदरो गजमुखः पाशदन्ताङ्कुशाभिः बिभ्रद्ध्येयो विघ्नहरः कामदस्तुरयाख्यं महागणपतये नमः। प्रार्थनां समर्पयामि। शङ्कारि चापशरभिन्नकरां त्वनेत्रां दिग्मेतरां चुकलया विलसत्किरीटां सिंहस्थितां ससुरसिद्धनतां च दुर्गां दूर्वानिभां दुरितवर्गहरां नमामि। प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणीं त्रैलोक्यवासिनामेड्ये लोकानां वरदा भव। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनं सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भये विस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते। दुर्गा महाकाली महालक्ष्मी महासरस्वत्यात्मकचण्डिका दुर्गान्तर्गतलक्ष्मीनरसिंहाय नमः। प्रार्थनां समर्पयामि। अग्निं प्रज्वलितं वन्दे जातवेदं हुताशनं सुवर्णवर्णमनलं समिद्धं विश्वतोमुखं यज्ञपुरुषाय नमः। प्रार्थनां समर्पयामि। कलशकीर्तिमायुश्च प्रज्ञा मेधां श्रियं भगं योग्यतां पापहानिं च पुण्यवृद्धिं च साधेत्। ಗಂಗಾ ಭಾಗೀರಥೆ ನಮಃ. ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ. ಯಜಮಾನ ವರ್ಗ ಇತ್ತೊಂದು ವಿಶೇಷವಾದ ಆ ಮಹಾಕಾಲಿ ಮಹಾಲಕ್ಷ್ಮಿ ಮಹಾಸರಸ್ವತಿ ಪನ್ಪಿನ ಮೂಜಿ ಸ್ವರೂಪಡು ಆ ಮಹಾತಾಯಿ ನಮ್ಮ ಸ್ವಸ್ತಿಕಾ ಮಧ್ಯಡು ಅಂಚನೆ ಮಂಡಲ ಮಧ್ಯಡು ಆವಾಹನೆ ಮಲ್ತೊಂದು ಯಥಾಶಕ್ತಿಯಾದ ಜಲಗಂಧ ಧೂಪದೀಪ ನೈವೇದ್ಯಾದಿ ಪಂಚೋಪಚಾರ ಪೂಜೆ ಧ್ಯಾನಾವಾಹನಾದಿ ಕಲ್ಪೋಕ್ತ ಧ್ಯಾನಾವಾಹನಾದಿ ಷೋಡಶೋಪಚಾರ ಪೂಜೆ ಮಾತ ಸಂದೀಕ ಮಲ್ತೊಂದು ನೈವೇದ್ಯ ಕಾಲಡು ಆ ಮಹಾತಾಯಿನ ಉದ್ದೇಶವಾದ ಆ ಸಪ್ತಶತಿ ಪಂಪಿನ 700 ಶ್ಲೋಕನಿ ನಮ್ಮ ಪಠನ ಮಲ್ತೊಂದು ಯಥಾಶಕ್ತಿಯಾದ ಆ ಪರಮಾನ್ನ ದ್ರವ್ಯನಿ ಆ ಆಹುತಿಯಾದ ಅಗ್ನಿ ಮಧ್ಯಡು ಕೊರ್ರೆಗುಲ್ಲ ಅವನಿ ಮಾತ ಮಹಾತಾಯಿ ಎಡ್ಡೆ ರೀತಿಯ ಮಾತ ಸ್ವೀಕಾರ ಮಾತ ಮಲ್ತೊಂದು ಮಹಾಕಾಲಿ ಸ್ವರೂಪಡು ನಂಗೆ ಬರ್ಪಿತ್ತಿಂಚಿ ದುರಿತ ದೋಷಳು ದೋ ಮಾತ ಇತ್ತಂಡಲ ಅವನಿ ಮಾತ ದೂರೀಕರಿಸೋಡು ಅಂಚನೆ ವಿಶೇಷವಾದ ಮಹಾಲಕ್ಷ್ಮಿ ಸ್ವರೂಪಡಿತ್ತೊಂದು ಎಡ್ಡೆ ರೀತಿಯ ಸಂಪತ್ತನ್ನು ನಂಗೆ ವಿಶೇಷವಾದ ಮಹಾತಾಯಿ ಅನುಗ್ರಹಿಸೋಡು ಅಂಚನೆ ಮಹಾ ಸರಸ್ವತಿ ಸ್ವರೂಪಡಿತ್ತೊಂದು ಎಡ್ಡೆ ರೀತಿಯ ಬುದ್ಧಿ ನಿಮಾತ ಪ್ರಚೋದನೆ ಮಲ್ಪಡು ಪಂಪಿನ ಒಂಜಿ ಎಡ್ಡೆ ರೀತಿಯ ಸಂಕಲ್ಪಂದಿಯೊಂದು ಈ ಸುಮುಹೂರ್ತೋಡು ಆ ಮಹಾತಾಯಿನ ಉದ್ದೇಶವಾದ ಆ ಪರಮಾನ್ನ ದ್ರವ್ಯ ನಿಮಾತ ದೇವರಿಗೆ ಆಹುತಿಯಾದ ಕೊರ್ರೆಗುಲ್ಲ ಐನಿ ಮಾತ ಮಹಾತಾಯಿ ಎಡ್ಡೆ ರೀತಿಯ ಸ್ವೀಕಾರ ಮಲ್ತೊಂದು ಐತ ಕಲ್ಪೋಕ್ತ ಫಲದಾನಿ ಮಾತ ಉಂಡು ಅವು ಪೂರ ಯಜಮಾನವರ್ಗಗೂ ಅಂಚನೆ ಈ ಗ್ರಾಮಗೂ ಸಂಬಂಧಪಟ್ಟಿನ ಮಾತ ಭಕ್ತವರ್ಗರಿಗೆ ಮಾತ ಅಗಲಗಳಿನ ಅಭೀಷ್ಟ ದಾನಿ ಮಾತ ಉಂಡು ಅತಿ ಶೀಘ್ರವಾದ ನೆರವೇರಿಸಾಕೊರ್ದು ಈ ಕ್ಷೇತ್ರ ಎಡ್ಡೆ ರೀತಿಡು ಬೆಳಗುಲಕ ಮಹಾತಾಯಿನ ಪರಿಪೂರ್ಣ ಅನುಗ್ರಹ ರಕ್ಷೆ ನಂಗೆ ಪ್ರಾಪ್ತಿ ಆವಡು ಬಂದು ಮಹಾಕಾಲಿ ಮಹಾಲಕ್ಷ್ಮಿ ಮಹಾಸ್ವರೂಪದಿ ಆಯಿತಿಂಚಿ ಆ ದುರ್ಗಾ ಮಹಾತಾಯಿಡ ಭಕ್ತಿಡ್ಲ ಶ್ರದ್ಧೆಡ್ಲ ಮಹಾತೈತ್ವನ್ ಪ್ರಾರ್ಥನೆ ಮಲ್ಪ ಮಹಾಕಾಲಿ ಮಹಾಲಕ್ಷ್ಮಿ ಮಹಾಸರಸ್ವತ್ಯಾತ್ಮಕ ಚಂಡಿಕಾ ದುರ್ಗಾಯ ನಮಃ. ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ. ನಮಸ್ಕರೋಮಿ. ನಮೋ ದೇವ್ಯೈ ಮಹಾದೇವ್ಯೈ ಶಿವಾಯಿ ಸತತಂ ನಮಃ. ನಮಃ ಪ್ರಕೃತೆ ಭದ್ರಾಯಿ ನಿಯತಾ ಪ್ರಣತಾ ಸ್ಮತಾಂ. ಓಂ ರಾತ್ರಿ ವ್ಯಕ್ಯದಾಯತೆ ರುದ್ರ ದೇವ್ಯಾ ಅರ್ಚಭಿಃ ವಿಶ್ವ ಅಧಿಶ್ವಾದಿತಾ ಓರ್ವಪ್ರ ಅಮರ್ತ್ಯ ನಿಮತೋ ದೇವ್ಯೋ ಉದ್ವತಾಃ ಜ್ಯೋತಿಷಾ ಬಾಧತೆ ತಮಾಃ ನಿರುತ್ಸಸಾರಮಸ್ಕೃತೋಷತಂ ದೇವ್ಯಾಯತೆ ಅಪೇದೋಹಾಸತೆ ತಮಾಃ सा नो अद्ययस्या वयं नितेयामन्न विक्महि वृक्षेण वासतिम्बयाः निग्रामासो अवीक्षत निबद्धन्तो निपक्षिणाः निश्चेना सश्चिदर्थिनाः यावया वृक्या अमृकं यवयस्ते नमोर्मे अथा नः सुतरा भव उपामापेऽपि च तव कृष्णं व्यक्तमस्थिता उषारणे वा यातया उपाते गा इवाकारं वृणीष्वदोहितर्दिवः रात्रिस्तमन्न जिग्गुषे। अस्य श्रीचण्डिका सप्तशतिका स्तोत्रमहामन्त्रस्य मार्कण्डेय ऋषि आद्या श्रीमहाकाली देवता अनुष्टुप् तृष्टुप् जगति पङ्क्तेश्छन्दांसि भुक्तिमुक्तिसिद्ध्यर्थे ओमे विनियोगः। अस्य श्रीचण्डिका सप्तशतिस्तोत्रमन्त्रप्रथमचरदस्य ब्रह्मा ऋषिः गायत्री छन्दः तमोगुणरूपिणी श्रीमहाकाली देवता नन्दाशक्तिः रक्तदन्तिका बीजम् ऐं कीलकम् अग्निस्तत्त्वं ऋग्वेदमूर्ति श्रीमहाकाली प्रसादसिद्ध्यर्थे ओमे विनियोगः। ॐ पादयो वाराख्यै नमः, नितम्बे नारसिंहे नमः, नाभौ चामुण्डाय नमः, कण्ठे माहेन्द्रे नमः, पृष्ठतो ब्रह्माण्ये नमः, दक्षिणभुजे वैष्णवे वामभुजे माहेश्वरी नमः, स्कन्धयो कौमार्ये नमः, मुखे कात्यायन्ये नमः, शिरसि शिवदूते नमः, हृदये शिवाय नमः, कुक्षो महाकाल भूमौ शाकम्बर्ये नमः, अन्तरिक्षे कौशिक्ये नमः, सर्वाङ्गे शिवाय नमः, स्वर्गे शमुतेजो जलज्वालामानि पावक्ये नमः। ॐ शमुतेजो जलज्वालामानि पावक्ये ॐ रां नन्दाय हृदयाय नमः। ॐ शमुतेजो ज्वलज्वालामानि पावक्ये ह्रीं रक्तदन्तिकाय हृदये स्वाहा। ॐ शमुतेजो ज्वलज्वालामानि पावक्ये रूं शाकम्बर्ये शिखायुष। ॐ शमुतेजो ज्वलज्वालामानि पावक्ये ह्रीं भीमाय कवचायुं। ॐ शमुतेजो ज्वलज्वालामानि पावक्ये रों भ्रामरे नेतत्रयाय षट्। शमुतेजो जलज्वालामानि पावक्ये रः चौदोदयस्राय वट। ॐ भूर्भुवस्सुरोमिति दिग्बन्धः। ॐ ह्रीं श्रीं हुं स्का प्रेम दश वक्त्रे दश भुजे दश पाते प्रभे त्रिंशल्लोचनमानी स्फुरद्दशनदंष्ट्रे भूमिरूपे तामसे योगनिद्रे हरिप्रबोधकारिणी मधुकैटनाशिनी चराचरवशीकरणि महामोहपटलविध्वंसिनी सर्वसौख्यप्रदे भगवति नमः स्वाहा। ॐ खड्गबाणगदाशूलशङ्खचक्रभुषुण्डिवृत परिगं कार्मुकं शीर्षं निश्चोदुदुरं ददो अमले कमलाले कदं त्वां स्तुतिभिस्तोसुमशक्तिज्ञां मधुकैटभजीवितान्तभूते शरणं मे भव शम्भुवल्लभे। खड्गं चक्रगदेशापरिगं बाणं शुण्डीं शिरः शङ्खं सन्दतीं करैस्त्रनेनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पादशिकां सेवे महाकालिकां यामस्तोत्वपिते हरो कमलजो हन्तं मधुं कैट। नमश्चण्डिका एवं जय त्वं देवी चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कालरात्रि नमो ॐ नमश्चण्डिकायै। ॐ तपस्यन्तं महात्मानं मार्कण्डेयं महामुनिं व्याचयच्व महातेजा जैवनि पर्यपृच्छता। ॐ ऐं मार्कण्डेय उवाच महाकाल्या इदन्न मम। ॐ सावर्णिसूर्यतनयो यो मनुकथ्यतेष्टमः निशामयतोत्पत्तिं विस्तरात् गतो मम स्व। ॐ महामायानुभावेन हितामन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवे स्व। ॐ स्वारोचिषेन्तरे पूर्वं चैत्रवं च समुद्भवः सुरतो नाम राजा भूः समस्ते क्षितिमण्डले। ॐ तस्य पालयते सम्यक् प्रजापुत्रा निमोरसान् बभूव शत्रो भूपाकोलाविद्युं चिनस्तदा। ॐ तस्य धैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनेऽर्पितैरुद्धे कोलाविद्युं च विर्जितः। ॐ ततः स्वपरमायान्तोऽन्तितदेशाधिपो भवत् आक्रान्तस्तमहाभागस्तैस्तदा प्रबलारिभिः। ॐ अमात्यैर्बलभिर्दुष्टैः दुर्बलस्ते दुरात्मभिः कोशो बलं चापरतं तत्रापि स्वप्रेतुतः। ॐ ततो मृगया व्याजेन हृतस्वाम्यस्य भूपतिः एकाकीयमारुह्य जगामगहनं वनम्। ॐ सतत्राश्वमद्राक्षी द्विजवर्यः समेन सह प्रशान्तश्वापदाकिरणं मुनिशिष्योपशोभितम्। ॐ तस्सौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे। ॐ सोचिन्तयत् तदा तत्र ममत्वा कृष्णमानसः। ॐ मत्पूर्वैः पालितं पूर्वं मया एनं पुरं विदत् मद्वृत्तैतैः सद्वृत्तैः धर्मतः पालते नमः। ॐ न जाने स प्रधानो मे शूरो हस्ते सदा मदः मम वीर्यविषं व्यातः कान्भोगानुपलप्स्यते। ॐ ये ममानुगता नित्यं प्रसादधनभोजनैः अनुरुत्यं द्रुवन्तेऽद्य कुर्वन्त्यन्यमहीभृताम्। ॐ असम्यग्वयशीलैस्ते कुर्वद्भिः सततं वयं सञ्चितस्सोति दुःखेन क्षयं कोशो गमिष्यति। ॐ एतच्चानिच्च सततं चिन्तयामास पार्थिवः तत्र विप्राचमाभ्याच वेषमेकं ददर्शसः। ॐ सपृष्ठस्तेन कस्तम्भो हेतुश्चात्र मनेन्द्रकः सचोकयो कस्मात् त्वं दुर्मना इव लक्ष्यते। ॐ इत्याकरणवचत्तस्य भूपते प्रणयोदितं प्रत्युवाच तं वैश्यप्रश्रयावनतो नृपम्। ॐ वैश्योवाच। ॐ समाधिर्नाम वैशोऽहमुत्पन्नो दीनाङ्कुले पुत्रधारै निरस्तश्च धनुलो बाधसाधुभिः। ॐ विहीनश्च धनीदारे पुत्रैराधाय मे धनं मनमभ्यागतो दुःखे निरस्तश्चाप्तबन्धुभिः। ॐ सोऽहं पुत्राणां कुचला कुचलात्मिकां प्रवृत्तिं सुजनानां च दाराणां चात्र संचितः। ॐ किन्नु तेषां गृहे क्षेमम् अक्षेमं किन्नु साम्प्रतम्। ॐ कथन्ते किन्नु सद्वृत्तादिवृत्ता किन्नु मे सुताः। ॐ राजोवाच। ॐ ईनिरस्तो भवालब्धे पुत्रदारादिभिर्धनैः। ॐ तेषु किं भवतः स्नेहम् अनुबध्नाति मानसम्। ॐ वैश्य उवाच। ॐ एवमेतद्यदा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरता मनः। ॐ यै सन्त्यज्यव्रतस्नेहं धनुलब्धि निराकृता पतिस्वजनहार्दं च हार्द्युते चैव मे मनः। ॐ किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रमणं चित्त्वं विगुणेष्वपि बन्धुषु। ॐ तेषां कृते मे निःश्वासो दुर्मनः सञ्चजायते। ॐ करोमि किं यन्न मनस्ते स्वप्रीतिषु निष्ठुरम्। ॐ मार्कण्डेय उवाच। ॐ ततस्थो सहितो विप्रतं मुनिं समुपस्थितौ। ॐ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः। ॐ कृत्वा ततो यथा न्यायं यतारं तेन संविदम् उपविष्टो कथा काञ्चिच्चक्रतुर्वैश्यपार्थिवौ। ॐ राजोवाच। ॐ भगवन् त्वामहं पृष्टमिच्छामेकं वदस्व तत्। ॐ दुःखायेन्मे मनसः स्वचित्तायत्यतां विना। ॐ मम त्वं गतराज्यस्य राज्याङ्गेषु क्लेशपि ज्ञानतोऽपि ताज्ञस्य किमेतन्मुनिसत्तमा। ॐ अयं च निकृतः पुत्रैदारे ततोचितः स्वजनेन च सन्त्यक्ष तेर्षु तथाप्यते। ॐ एवमेष तदाहं च द्वावप्यत्यन्तदुःखितो दुष्टदोषेऽपि विषये मम त्वा कृष्णमानसो। ॐ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्ते च भवत्येषा विवेकान्तस्य मूढता। ॐ ऋषिरुवाच। ॐ ज्ञानमस्ति तमस्तस्ति जन्तोर्विषयगोचरे विषयाश्च महाभाग यान्ति चैवं पृथक् पृथक्। ॐ दिवान्धा प्राणिनः केचिद्रात्रावन्धास्तापरे केचिद्दिवाता रात्रौ प्राणिनस्तुल्यदृष्टयः। ॐ ज्ञानिनो मनुजा सत्यं किन्नु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः। ॐ जानन्त तन्मनुष्याणामित्येषां मृगपक्षिणां मनुष्याणां च इत्येषां तुल्यमन्यस्ततो भयोः। ॐ ज्ञानेऽपि सति पश्यैतां पतङ्गां च वचञ्चुषो क्षणमोक्षात्रतान्मोहा पीड्यमाना न भिक्षुता। ॐ मानुषा मनुषव्या प्रसन्ना वरदा नृणां भवति मुक्तये। ॐ सा विद्या परमा मुक्तिर्हेतुभूता सनातनी। ॐ संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। ॐ राजोवाच। ॐ भगवन् का सा देवी महामायेत्यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्य च किं द्विजा। ಓಂ ಯತ್ಪ್ರಭಾವಾ ಚ ಸಾ ದೇವಿ ಯತ್ಸ್ವರೂಪ ಇದುದ್ಭವಾ ಓಂ ತತ್ಸರ್ವಂ ಶ್ರೋತುಮಿಚ್ಛಾಮಿ ತತ್ವ ಬ್ರಹ್ಮವಿದಾಂಬರ. ಓಂ ಋಷಿರುವಾಚ. ಓಂ ನಿತ್ಯೈವ ಸಾ ಜಗನ್ಮೂರ್ತಿಸ್ತಯಾ ಸರ್ವಮಿದಂ ತತಂ. ಓಂ ತಥಾಪಿ ತತ್ತಮೋತ್ಪತ್ತಿರ್ಬಹುಧಾ ಶ್ರೂಯತಾಂ ಮಮ. ಓಂ ದೇವಾನಾಂ ಕಾರ್ಯಸಿದ್ಧ್ಯರ್ಥಂ ಆವಿರ್ಭವತಿ ಸಾ ಯದಾ ಉತ್ಪನ್ನೇತಿ ತದಾ ಲೋಕೆ ಸಾ ನಿತ್ಯಾಪಿ ವಿಧೀಯತೆ. ಓಂ ಯೋಗನಿದ್ರಾಮಿದಾ ವಿಷ್ಣುರ್ಜಗತ್ತೆ ಕಾರಣಮೀಕೃತೆ ಆಸ್ತೀರೇಶಮುಜತ್ಕಲ್ಪಾಂತೆ ಭಗವಾನ್ ಪ್ರಭೋ. ಓಂ ತದಾ ದ್ವಾವಸುರೋ ಘೋರೋ ವಿಖ್ಯಾತೋ ಮಧುಕೈಟಭೋ ವಿಷ್ಣುಕರ್ಣಮಲೋದ್ಭೂತೋ ಹಂತುಂ ಬ್ರಹ್ಮಾಣಮುದ್ಯತೋ. ಓಂ ಸನಾಭಿಕಮಲೆ ವಿಷ್ಣೋತಿತೋ ಬ್ರಹ್ಮ ಪ್ರಜಾಪತಿಃ ತುಷ್ಟ್ವಾ ತ್ವಾವಸುರೋ ಚೋಗ್ರೋ ಪ್ರಸುಪ್ತಂ ಚ ಜನಾರ್ದನಂ. ಓಂ ತುಷ್ಟಾವಯೋಗನಿದ್ರಾಂತಾಂ ಏಕಾಗ್ರತಯಸ್ಥಿತಃ ವಿಭೋಜನಾರ್ಥಾಯ ಹರಿರ್ಹರಿನೇತ್ರಕೃತಾಲಯಾಂ. ಓಂ ವಿಶ್ವೇಶ್ವರೀಂ ಜಗದ್ದಾತ್ರೀಂ ತಿಥಿಸಂಹಾರಕಾರಿಣೀಂ ನಿದ್ರಾಂ ಭಗವತೀಂ ವಿಷ್ಣೋರ್ತುಲಾಂ ತೇಜಸಪ್ರಭೋ. ಓಂ ಬ್ರಹ್ಮೋವಾಚ. ಓಂ ತುಂ ಸ್ವಾಹ ತುಂ ಸುಧಾ ಸಂಮೇವ ಷಟ್ಕಾರಸ್ವರಾತ್ಮಿಕಾ ಸುಧಾ ತುಮಕ್ಷರೇ ನಿತ್ಯೇ ತ್ರಿತಾ ಮಾತ್ರಾತ್ಮಿಕಾ ಸ್ಥಿತಾ. ಓಂ ಅರ್ಧಮಾತ್ರಾ ಸ್ಥಿತಾ ನಿತ್ಯಾ ಯಾನುಚ್ಚಾರ್ಯ ವಿಶೇಷತಃ ತುಮೇವ ಸಂಧ್ಯಾ ಸಾವಿತ್ರಿ ತ್ವಂ ದೇವಿ ಜನನೀ ಪರಾ. ಓಂ ತ್ವಯೇ ತದ್ದಾರಿತೆ ವಿಶ್ವಂ ತೇ ತತ್ತಜ್ಜತೆ ಜಗತೋ ತ್ವಯೇ ತತ್ಪಾಲತೆ ದೇವಿ ತ್ವಮತ್ಯಂ ತೇಜ ಸರ್ವದಾ. ಓಂ ಸೃಷ್ಟೌ ಸೃಷ್ಟಿರೂಪಾ ತ್ವಂ ತಿಥಿರೂಪಾ ಚ ಪಾಲನೆ ತಥಾ ಸಂಹೃತಿರೂಪಾಂತೆ ಜಗತೋಸ್ಯ ಜಗನ್ಮಯೇ. ಓಂ ಮಹಾಮುದ್ಯಾ ಮಹಾಮಾಯಾ ಮಹಾಮೇಧಾ ಮಹಾಸ್ಮೃತಿ ಮಹಾಮೋಹಾ ಚ ಭವತಿ ಮಹಾದೇವಿ ಮಹೇಶ್ವರಿ. ಓಂ ಪ್ರಕೃತಿಸ್ತ್ವಂಚ ಸರ್ವಸ್ಯ ಗುಣತ್ರಯ ವಿಭಾವಿನಿ ಕಾಲರಾತ್ರಿರ್ಮಹಾರಾತ್ರಿರ್ಮೋಹರಾತ್ರಿಶ್ಚ ದಾರುಣಾ. ಓಂ ತ್ವಂ ಶ್ರೀ ತ್ವಮೇಶ್ವರಿ ತ್ವಂ ಹ್ರೀ ತ್ವಂ ಬುದ್ಧಿರ್ಬೋಧಲಕ್ಷಣಾ ಲಜ್ಜಾ ಪುಷ್ಟಿಸ್ತಥಾ ತುಷ್ಟಿಸ್ತ್ವಂ ಶಾಂತಿಃ ಶಾಂತಿರೇವ ಚ. ಓಂ ಖಡ್ಗಿನಿ ಶೂಲಿನಿ ಘೋರಾ ಗದಿನಿ ಚಕ್ರಿಣಿ ತಥಾ ಶಂಕಿನಿ ಚಾಪಿನಿ ಬಾಣಭುಷುಂಡಿ ಪರಿಗಾಯುಧಾ. ಓಂ ಸೌಮ್ಯಾ ಸೌಮ್ಯತರಾಶೇಷ ಸೌಮ್ಯಭ್ಯವಸ್ತುಂದರಿ ಪರಾಪರಾಣ ಪರಮಾ ತ್ವಮೇವ ಪರಮೇಶ್ವರಿ. ಓಂ ಯಚ್ಚ ಕಿಂಚಿತ್ ಕ್ವಚಿದ್ವಸ್ತು ತದ್ವಾಖಿಲಾತ್ಮಿಕೆ ತತ್ ಸರ್ವಸ್ಯ ಯಾ ಶಕ್ತಿಃ ಸಾ ತ್ವಂ ಕಿಂ ಸೂಯಸೇ ಮಯಾ. ಓಂ ಯಯಾ ತ್ವಯಾ ಜಗತ್ಸೃಷ್ಟಾ ಜಗತ್ಪಾತತ್ಯೋ ಜಗತ್ ಸೋಪಿ ನಿದ್ರಾವಶಂ ನೀತಃಕಸ್ತ್ವಾಂ ತೋತುಮಹೇಶ್ವರಃ. ಓಂ ವಿಷ್ಣುಶರೀರಗ್ರಹಣಮಹಮೀಶಾನ ಏವ ಚ ಕಾರಿತಾಸ್ತೆ ತೋತಸ್ತ್ವಾಂ ಕಸ್ತೋತುಂ ಶಕ್ತಿಮಾನ್ ಭವೇತ್. ಓಂ ಸಾತ್ವಮಿತ್ವಂ ಪ್ರಭಾವೈ ಸ್ವೈ ಉದಾರೇ ದೇವಿ ಸಂಸುತಾ ಮೋಹಿತೋ ದುರಾದರ್ಶೋ ಸುರೋ ಮಧುಕೈಟಭೋ. ಓಂ ಪ್ರಬೋಧಂಚ ಜಗತ್ಸ್ವಾಮಿ ನಿಯತಾ ಮಚ್ಯುತೋ ಲಘು. ಓಂ ಬೋಧಶ್ಚಕ್ರೇತಾಮಸ್ಯ ಹಂತು ಮೇ ತೋ ಮಹಾಸುರೌ. ಓಂ ಋಷಿರುವಾಚ. ಓಂ ಏವಂ ಸ್ತುತಾ ತಥಾ ದೇವಿ ತಾಮಸಿ ತತ್ರ ವೇದಸಾ ವಿಷ್ಣೋ ಪ್ರಬೋಧನಾರ್ಥಾಯ ನಿಹಂತುಂ ಮಧುಕೈಟಭೋ. ಓಂ ನೇತ್ರಾಸಿನಾಸಿಕಾ ಬಾಹುಹೃದಯೇಭ್ಯಸ್ತತೋರ್ಸಾ ನಿರ್ಗಮ್ಯ ದರ್ಶನೆ ತಸ್ಥೋ ಬ್ರಹ್ಮಣೋ ವ್ಯಕ್ತಜನ್ಮನಃ. ಓಂ ಉತ್ತಸ್ಥೌತ ಜಗನ್ನಾಥಸ್ತಯಾ ಮುಕ್ತೋ ಜನಾರ್ದನ ಏಕಾರಣವೇಶೈನ ತತಸ್ಸ ದರ್ಶೇಚಿತೋ. ಓಂ ಮಧುಕೈಟಭೋ ದುರಾತ್ಮಾನೋ ಮತಿವೀರ್ಯಪರಾಕ್ರಮೋ ಕ್ರೋಧರಕ್ತೇಕ್ಷಣಾವತ್ವಂ ಬ್ರಹ್ಮಾಣಂ ಜನಿತೋದ್ಯಮೋ. ಓಂ ಸಮುತ್ಥಾಯ ತತಸ್ತಾಭ್ಯಾಂ ಯುಧೆ ಭಗವಾನ್ ಹರಿಃ ಪಂಚವರ್ಷತಹಸ್ರಾಣಿ ಬಾಹುಪ್ರಹರಣೋ ವಿಭೋ. ಓಂ ತಾವಪ್ಯತಿಬಲೋನ್ಮತ್ತೋ ಮಹಾಮಾಯಾ ವಿಮೋಹಿತೌ. ಓಂ ಉಕ್ತವಂತೋ ವರೋಸ್ಮತ್ತೋ ವ್ರಿಯತಾಮಿತಿ ಕೇಶವಂ. ಓಂ ಶ್ರೀ ಭಗವಾನುವಾಚ. ಓಂ ಭವೇತಾಮತಿ ಮೇ ತುಷ್ಟೋ ಮಮ ಮಧ್ಯ ಉಭಾವಪಿ. ಓಂ ಕಿಮನ್ನೇನ ವರಿಣಾ ತ್ರಯೇತಾವೃದ್ಧಿವೃतं ಮಯಾ. ಓಂ ಋಷಿರುವಾಚ. ಓಂ ವಂಚಿತಾಭ್ಯಾಮಿತಿ ತದಾ ಸರ್ವಮಾಪೋಮಯಂ ಜಗತ್ ವಿಲೋಕಿತಾಭ್ಯಾಂ ಗತಿತೋ ಭಗವಾನ್ ಕಮಲೇಶಣಃ. ಓಂ ಆವಾಂ ಜಹಿ ನೇತ್ರೋರ್ವಿ ಸಲಿಲೇನ ಪರಿಪ್ಲುತಾ. ಓಂ ಋಷಿರುವಾಚ. ಓಂ ತತೆ ತಿಕ್ತ್ವಾ ಭಗವತಾ ಶಂಖಚಕ್ರಗದಾವೃತಾ ಕೃತ್ವಾ ಚಕ್ರೇಣ ವೈಛಿನ್ಯ ಜಗನೇ ಶಿರಸೀತಯೋಃ. ಓಂ ಏವಮೇಷಾ ಸಮತ್ಪನ್ನ ಬ್ರಹ್ಮಣಾ ಸಂಸ್ತುತಾ ಸ್ವಯಂ ಪ್ರಭಾವಮಸ್ಯ ದೇವ್ಯಾಸ್ತು ಭೂಯಃ ಶೃಣು ವದಾಮಿ ತೇ ಐಂ ಓಂ ಸ್ವ. ಸ್ವಸ್ತಿ ಶ್ರೀ ಮಾರ್ಕಂಡೇಯ ಪುರಾಣೇ ಸಾರ್ಣಿಕೆ ಮನ್ವಂತರೇ ದೇವಿ ಮಹಾತ್ಮೆ ಪ್ರಥಮಃ ಜಗದಂಬಾರ್ಪಣಮಸ್ತು. ನಮೋ ದೇವ್ಯೈ ಮಹಾದೇವ್ಯೈ ಶಿವಾಯೈ ಸತತಂ ನಮಃ. ನಮಃ ಪ್ರಕೃತಿ ಭದ್ರಾಯೈ ನಿಯತಾ ಪ್ರಣತಾಸ್ಮತಾ. ಆಪದಂ ಮೇ ನಾಶಯ ನಾಶಯ ಸಂಪದಂ ಮೇ ಪ್ರಾಪಯ ಪ್ರಾಪಯ. ಸಕಲಮನೋರಥಾಂ ಸಾಧಯ ಸಾಧಯ. ದುರ್ಗಾಂ ದೇವೀಂ ಶರಣಮಹಂ ಪ್ರಪದ್ಯೆ. ಮಹಾಕಾಳ್ಯೈ ನಮಃ. ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ. ಅಸ್ಯ ಶ್ರೀ ಚಂಡಿಕಾ ಸಪ್ತಶತಿ ಸ್ತೋತ್ರ ಮಂತ್ರ ಮಧ್ಯಮಚರತಸ್ಯ ವಿಷ್ಣುಋಷಿಃ ವಿಷ್ಣುಚ್ಛಂದ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮೀರ್ದೇವತಾ ರಜೋಗುಣರೂಪಿಣಿ ಶಾಕಂಬರಿ ಶಕ್ತಿ ದುರ್ಗಾ ಬೀಜಂ ಹ್ರೀಂ ಕೀಲಕಂ ವಾಯುಸ್ತತ್ವಂ ಯಜುರ್ವೇದಮೂರ್ತಿ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮೀ ಪ್ರಸಾದ ಸಿದ್ಧ್ಯರ್ಥೇ ಓಮೇ ವಿನಿಯೋಗ. ಪಾದಯೋ ವಾರಾಖ್ಯೈ ನಮಃ. ನಿತಂಬೇ ನಾರಸಿಂಹೇ ನಮಃ. ನಾಭೌ ಚಾಮುಂಡಾಯ ನಮಃ. ಕಂಠೇ ಮಾಹೇಂದ್ರೇ ನಮಃ. ಪೃಷ್ಠತೋ ಬ್ರಹ್ಮಾಂಡೇ ನಮಃ. ದಕ್ಷಿಣವಿಜಯ ವೈಷ್ಣವೇ ನಮಃ. ವಾಮುಜೇ ಮಾಹೇಶ್ವರೇ ನಮಃ. ಸ್ಕಂದಯೋ ಕೌಮಾರೇ ನಮಃ. ಮುಖೇ ಕಾತ್ಯಾಯನೇ ನಮಃ. ಶಿರಸೇ ಚತುರ್ಥೇ ನಮಃ. ಹೃದಯೇ ಶಿವಾಯ ನಮಃ. ಕುಕ್ಷೋ ಮಹಾಕ ಭೂಮೌ ಶಾಕಂಬರೀ ನಮಃ. ಅಂತರಿಕ್ಷೇ ಕೌಶಿಕ್ಯೇ ನಮಃ. ಸರ್ವಾಂಗೇ ಶಿವಾಯ ನಮಃ. ಸ್ವರ್ಗೇ ಶಂಭುತೇಜೋ ಜಲಜ್ವಾಲಮಾನಿಪಾವಕ್ಯೇ ಓಂ ಶಂಭುತೇಜೋ ಜಲಜ್ವಾಲಮಾನಿಪಾವಕಿ ರಾಮ್ ನಂದಾಯ ಹೃದಯಾಯ ನಮಃ. ಓಂ ಶಂಭುತೇಜೋ ಜಲಜ್ವಾಲಮಾನಿಪಾವಕಿ ರೀಂ ರಕ್ತಂತಿಕಾಯ ಹೃದಯ ಸ್ವಾಹ. ಶಂಭುತೇಜೋ ಜಲಜ್ವಾಲಮಾನಿಪಾವಕಿ ರೂಂ ಶಾಕಂಬರಿ ಶಿಖಾವಿಷ. ಶಂಭುತೇಜೋ ಜಲಜ್ವಾಲಮಾನಿಪಾವಕಿ ರೈಂ ಭೀಮಾಯ ಗೋಚಾಯ ಹುಂ. ओम शमुतेजो जलज्वालामानिपावकीर ओम भ्रामरी नितत्रयाय औषट ओम शमुतेजो जलज्वालामानिपावकीर हरज्योतिस्राय पट ओम अष्टादशवक्त्रेष्टादशभुजेष्टादशपादेन प्रभे चतुःपञ्चाशल्लोचनमालिनी महालक्ष्मीराजितमहिषासुरसेनानि महिषासुरमर्दिनी सकलैश्वर्यसिद्धिकरि महामोहपटलविध्वंसिनी सर्वलोक्यप्रदे भगवति नमः स्वाहा। ओम सर्वदेवशरीरेभ्यो हैर्भूतामितप्रभा त्रिगुणा सा महालक्ष्मी साक्षान् महिषमर्दिनी श्वेतानानितभुजश्वेतस्तनमण्डला रक्तमध्या रक्तपादा निधिजङ्गोरुन्मदा सुवृत्तजगना चत्रमाल्याम्बरविभूषणा त्रासुलेपना कान्तिरूपसौभाग्यशालिनी अष्टादशभुजाभुजसहस्राभुजा सती आयुधान्यत्र वक्ष्यन्ते दक्षिणादकरक्रमात् अक्षमालाशकमलं काणाशकुशं गदा चक्रं त्रिशूलं परशुशङ्खघण्टेशपाशकः शक्तिदण्डो चर्मपात्रं पानपात्रं कमण्डलो अलङ्कृतभुजामेऽपि आयुधे कमलासनां सर्वदेवमयीमीशा महालक्ष्मीमां नृपा पूजे सर्वलोकानां सदेवानां प्रभुर्भवेत् परमागतिरम्बिके मयेमो चरणौ ते महिषासुरारिणौ सुरलोकसमस्तवन्दनीयो सुचितं सुचेतसाम्। ॐ रां ह्रीं श्रीं क्लीं सर्वजनमोहिनी चण्डिकायै नमः। ॐ नमः चण्डिकायै। ॐ जय त्वं देवी चामुण्डे जय भूतापहारिणि जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। ॐ अक्षसृक्परशुं गदेषु कुसुमं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलं घण्टां सुराभाजनं शूलं पाशसुदर्शिनेषु हस्ते प्रसन्नानां सेवे सैर्भमर्दिनीं महालक्ष्मीं सरोजस्थितां महालक्ष्मी नमः। ॐ ह्रीं ऋषुर्वाच स्वा महालक्ष्म्या इदं नमः। ॐ देवासुरमवद्युद्धं पूर्णमदशतं पुरा महिषेतुराणामधिपे देवानां च पुरन्दरे। ॐ तत्रासुरैर्महावीरे देवसैनं पराजितं जित्वा सकला देवानिन्द्रोऽभून्महिषासुरः। ॐ ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य कदा तत्रेत्रेश गरुडध्वजो। ॐ यथा वृत्तं तयो तद्दन्महिषासुरचेटितं ततया कथयामासुर्देवापि भुविस्तरम्। ॐ सूर्येन्द्रयाज्ञनिलेन्दूनायमस्य वरुणस्य चान्ये चां चाधिकारां तत्त्वयमेवाधितिष्ठति। ॐ स्वर्गा निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। ॐ एतद्वक्कदितं सर्वम् अमरारिवचेटितं चरणं च प्रबन्धात्मा वदत्तस्य विचिन्त्यताम्। ॐ इत्थं निशम्य देवानां चांसि मधुसूदना चकारकोपं शम्भुश्च प्रकुटीकुटिलाननो। ॐ ततोऽधिको पूर्णस्य चक्रिणो मिथुनात्तथा निश्चक्रा महत्तेजो ब्रह्मणः शङ्करस्य च। अन्येषां चैव देवानां चक्रादीनां शरीरतः निर्गतन्तु महत्ये तच्चैकं समगच्छत। ॐ अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरा तत्र ज्वाला व्याप्तदिगन्धरम्। ॐ अतुलं तत्र तेजः सर्वदेवशरीरजम् एकस्तब्धतमोन्नारिव्याप्तलोकत्रयं तुषा। ओमिदभूच्छाम्भवं ते दत्तेन जाजितं मुखं यामेन चाभवन् केशबाहो विष्णुतैजसा। ॐ सौमेन स्तनयोरुग्मं मध्यं चैन्द्रेण चाभवतो वारुणे तुजङ्गोरो नितम्बस्तेजसा भवः। ॐ ब्रह्मणस्तेजसा पादौ तदङ्गुर्लोकतेजसा वसूनां च कराङ्गुल्यकौबेरेणे च नासिका। ॐ तस्या तु दन्ता सम्भूता प्राजापत्येन तेजसा नयनत्रतयं जज्ञे तथा पावकतेजसा। ॐ प्रवोचु सन्ध्योच्चेदश्रवणामनिलस्य च अन्येषां चैव देवानां सम्भवतेषां च वा। ॐ ततः समस्तदेवानां तेजोराशिसमुद्भवां तामिलोकेमिदं प्राभुवमरा महिषार्जिताः। ॐ ततो देवा तदुत्तस्यै स्वान्य स्वान्यायुधानि च शूलं शूलाद्विनुत्कृष्य ततो तस्यैपि नागदृक्। ॐ चक्रं च दत्तवान् कृष्णः संस्फाटित चक्रतः शङ्खं च वरुणशक्तिं ददौ तस्यै हुताशनः। ॐ मारुतो दत्तवां चापं बाणपूर्णे तते च ते वज्रवेन्द्रसमुत्पाटिकुलशादमराधिपः। ॐ ददौ तस्यै सहस्राशो घण्टामैर्वदात् गजात् कालदण्डादमोदण्डं पाशं चामुपतिर्ददौ। ॐ प्रजापतिचाक्षमालां दतो ब्रह्माकमण्डलं समस्तरोमकोपेशुरश्मीं दिवाकरः। ॐ कालश्च दत्तवान् खड्गं तस्यै चर्म च निर्मलं क्षीरोदश्चामलं हारं अजरे तथाम्रे। ॐ चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरां सर्वबाहुषु। ॐ नूपुरो विमलो तद्वद्ग्रैवैकमनुत्तमम् अङ्गुलीकरत्नानि समस्ता सुङ्गुलीषु च। ॐ विश्वकर्मा ततो तस्यै परशुं चातिनिर्मलं वस्त्राणि नैकरूपाणि तथा भेद्यं च तं च तम्। ॐ अम्लानपङ्कजामालां चिरस्सुरचिजापराम् अददस्तस्यै पङ्कजं चातिशोभनम्। ॐ हिमवान् वां सिंहं रत्नानि विविधानि च ददावशूनिं सुरयापानपात्रं तनाधिपः। ॐ शेषच्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै दत्ते प्रतिवीमाम्। ॐ अन्यैरपि सूर्यैर्देवी भूषणे आयुधैस्तथा सम्मानि च नादोचै चाट्टा सम्मुहुर्मुहुः। ॐ तस्या नादेन घोरेण कृत्तमामूरितं तपः अमायतातिमहता प्रतिशब्दो महानभूत्। ॐ चक्षुः सकला लोका समुद्रा च जगम्भिरे चचालवसुधा चेलुः सकला च महीधरा। ॐ जयेति जैवाचमुजा तामोच सिंहवाहिनीं तुष्टवर्मनये चैनां भक्तिनम्रात्ममूर्तयः। ॐ दृष्ट्वा समत्तं संक्षुब्धं त्रैलोक्यमरारयः सन्नद्धा किल सैन्यास्ते समत्तत्तुरुदायुधाः। ओम आख्यमेतदिति क्रोधाताभाष महिषासुराभ्यधावततं शब्दं शैशेरसुरैरुतः। ओम सतदर्शोतो देवीं व्याप्य लोकत्रयां च पाताक्रान्त्याद्भवं किरीटो लिखितामराम्। ओम शोभिता शेषपातालां धनुर्जानिस्सुनीतां दिशोपयुतहस्त्रेण समन्ताद्व्याप्य संचिताम्। ओम ततः प्रवृत्ते युध्यं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्ति आदिपितदिगन्तरम्। ओम महिषासुरसेनानि चक्षुराख्यो महासुरायुधे चामरश्चानि चतुरङ्गबलान्वितः। ओम रतानामयुते षड्विरोधग्राख्यो महासुरा अयुध्यतायुतानां च सहस्रेण महानो। ओम पञ्चाशद्भिश्चनियुते असुलो महासुरा अयुतानां शते षड्भिर्भास्कलो युधेरणे। ओम गजवाजसहस्रौघै अनेकै परिवारिता वृतो रतानां कुट्या च युध्यादस्मिन्न युध्यता। ओम बिडालाख्यो युतानां च पञ्चाशद्भिरतायुधे युधे संयुगे तत्र रतानां परिवारितः। ओम अन्ये च तत्रायुतशो रतनागहिरुतायुधसंयुगे देव्या सह तत्र महासुराः। ओम कोटिकोटिसहस्रैतुरतानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः। ओम तोमरै बिन्दिबालै च शक्तिभिर्मुसलैस्तथा युधसंयुगे देव्या खड्गैः परशुभट्टिशैः। ओम केचिच्च चक्षुशक्तिः केचित् पाशां च ताम्रे देवीं खड्गप्रहारैः स्तुतेतां मन्तुं प्रचक्रमः। ओम सापि देवी ततस्तानि शस्त्राणि चण्डिका लीलयो प्रचिच्छेद यत्रात्र वर्षिणी। ओम अनायास्ताना देवी स्तूयमाना सुदर्शमे ममोचात्रदेहे च यत्राण्यत्राणि चेश्वरी। ओम सोऽपि क्रुद्धो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेषु हुताशनः। ओम निःश्वासां विमुचेयां च युध्यमाना रणेमिका तयैव सद्यः सम्भूता गणा च सहस्रशः। ओम योधिस्ते परशुभिर्बिन्दिबालासि पट्टिशै नाशयन्तो सुरगणां देवी शक्तिप्रब्रह्मिता। ओम अवादयन्तपटहान् गणाशङ्कां च ताम्रे मृदङ्गाच तथैवान्ये तस्मिन् युद्धमहोत्सवे। ओम ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजगान महासुरान्। ओम पातयामास चैवान्यान् घण्टासनोमोहितान् असुरान् विभाषेण बद्ध्वा चान्यान् कर्षयत्। ओम केचिद्विधा कृतातीष्णैः खड्गपातैः तथा पदैः विपोतिता निपातेन गदया भविषीरते। ओम विमुश्च केचिद्रुदरं मुसलेन वृषं हताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्यते। ओम निरन्तराचरोगेण कृता केचिद्रणाजरे सेनानुकारेण प्राणान् मम शस्त्रदशार्दनाः। ओम केषां चिद्भावश्चिन्नश्चिन्नग्रीवासता परे शिरांसि पेतुरन्ये चामन्ये मध्ये विदारिताः। ओम विच्छिन्नजङ्गास्तु परे पेतुरुर्व्यामहासुरा एकबाहुभक्तिकरणा केचिद्देव्यादिता कृताः। ओम छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिता अनुतश्चा परे तत्र उद्येतुरिलयाशिताः। ओम कबन्धा छिन्नशिरसा दृष्टिपाणया दृष्टदृष्टेति वाचन्तो देवी मन्ये महासुराः। ओम पातितैरतनागाश्वै असुरैष वसुन्धरा अगम्याता भवत्तत्र यत्र भूसमहारणः। ओम शोणितो गामहानद्यः सद्यस्तत्र पुतस्रवो मध्ये चासुरैन्यस्य वाराणां सुरवाजिनाम्। ओम क्षणेन तन्महासैन्यम् असुराणां चतामिकान्यनेक्षयं यतावन्यतृणदारु महाचयम्। ओम स च सिंहो महानादं मुस्तृजन्तुतकेसरा शरीरेभ्यो मरारीणां सुनिचिन्वति। ओम देव्या गणेशदै तत्र कृतं युद्धं तथासुरैः एतेषां चतुषुर्देवा पुष्पवृष्टिमुचो दिवि। स्वस्ति श्रीमार्कण्डेयपुराणे सारणके मन्वन्तरे देवी माहात्म्ये द्वितीयः। ओम नमो देव्यै महादेवी शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मता। ओम उद्यद्भानुसहस्रकान्तिमरुणक्षोमा शिरोमालिकां रक्तालिप्तपयोधरां जोमटैं विद्यामपीतिं वरं हस्ताब्जै ददतीं त्रिनेत्रविदुवक्तारविन्दश्रियं देवीं बद्धहिमां चुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ओम ऋषिर्वाच। ओम निहन्नमानं तस्यै नमः लोके महासुरां सेनानि चक्षुरकोपादेयोद्मतामिकाम्। ओम सदेवीं चरवर्षेण मवर्चसमरेसुरः यथा मेरुगृहे तोयवर्षेण तोयोदः। ओम तस्य चित्वा तो देवी लीलैव शरोत्करां जगान् स्वर्गान् बाणैरिन्तारं चैव वाजिनाम्। ओम चिच्चेदसद्योदुं चातिसमिश्रितं विव्याध चैव गात्रेषु छिन्नतन्वा नमाशुकैः। ओम सचिन्नतन्वा विरतो हताशो हतसारथिः अभ्यधावचतां देवीं खड्गजर्मधरोऽसुरः। ओम सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनीम् आजगामभुजे सव्ये देवीमप्यतिवेगवान्। ओम तस्या खड्गोभुजं प्राप्य नृपनन्दना ततो जग्राशूलं सकोपादरुणलोचनः। ओम चिक्षेपयतस्तु भद्रकाल्या महासुरा जाज्वल्यमानं तेजोभिरविमामरात्। ओम दृष्ट्वा तथा तच्चूलं देवी शूलमुञ्चता तेन तच्च निधानीतं शूलं च महासुरः। ओम हते तस्मिन् महावीरे महिषस्य समोपतो आजगामगजारूढच्चामरत्रदशार्दनः। ओम सोऽपि शक्तिमुमोचास्त देव्या तामम्बिका द्रुतं हुङ्काराभ्यता भूमौ पातयामास निष्प्रभाम्। ओम भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्विता चिक्षेपचामरशूलं बाणैः सुदृशाच्चिनत्। ओम ततः सिंहसमुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधेतेनो चैतदचारिणा। ओम युध्यमानो ततस्तौ तस्मानागामहीं गतो यूदाति संरब्धौ प्रहारैरतिदारुणैः। ततो केव्यात्कमुत्पत्ति च मृगारिणाकारप्रहारिणे शिरश्चामरस्य पृथक्कृतम् ॐ उदग्रस्य रणे देव्याशला वृक्षादिबृहतः दन्तमुष्टितले चैव करालश्च निपातितः ॐ देवी क्रुद्धा गदापाते चूर्णयामास चोदतं बाष्कलं विन्निपाणेन पाणिताम्रं ततान्तकम् ॐ उग्रास्य मुग्रवीरेण च तथैव च महानुं त्रिनेत्रा चतुर्शूलेन जगान परमेश्वरी ॐ बिडालास्यासिनाकायात् पातयामास विशिरा दुर्धरं दुर्मुखो चोभो शरीर्निर्णयमक्षयम् ॐ एवं संक्षीयमाणे दुसैने महिषासुरः माहिषेण स्वरूपेण त्रासयामास ताङ्गणान् ॐ काञ्चित्तुण्डपरारेण कुरक्षेपे तथा परां लाङ्गूलदाटितां चान्यां शृङ्गाभ्यां च विदारितान् ॐ वेगेन काञ्चितपरान्नादेन भ्रूणेन च निःश्वासपोनेनान्यां पातयामास भूतले ॐ निपात्य प्रमतानीकमभ्यधावत सोऽसुरः सिंहं मन्तुं महादेव्या कोपं चक्रे ततोमिका ॐ सोऽपि कोपान् महावीरः कुरक्षुण्णमहीतला शृङ्गाभ्यां पर्वतां निच्चां चिक्षेपत्रिनाद च ॐ वेगभ्रमणविक्षुण्णा महीतस्य विशीरिता लाङ्गुलेन तश्चाब्धिप्लावयामास सर्वतः ॐ द्रुतशृङ्गविभिन्ना सखण्डं खण्डं योर्गना श्वासा निलास्ता शतशो निवेतुर्नभसोचला ॐ इति क्रोधसमाद्वातुमापतन्तुं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वदाय तदा करोत् ॐ सा क्षिप्त्वा तस्य वैपाशं तं बबन्ध महासुरं तत्याजमायुषं रूपं सोऽपि महामृदे ॐ ततः भवः सद्यो यावत्यस्यामिकार्षः चिरन्त्यतात्पुरुषः खड्गपाणिरदर्शता ॐ तथैवाशुपुरुषं जीवी चिच्चेदसायके तं खड्गचर्मणा सार्धं ततसो महागज ॐ सिंहं तं जगर्ष जगर्षदा कर्षदस्तुकरं देवी खड्गेन निरगृन्तता ॐ ततो महासुरो भूयो माहिषम् उपरातिता तथैव क्षोभयामास त्रैलोक्यं तचराचरम् ॐ ततः क्रुद्धा जगन्माता चण्डिका पादमुत्तमं भवौ पुनः पुनः चैव जहाचारुणलोचना ॐ ननर्दचातुरस्वपि बलवीर्यमतोद्यता विषाणाभ्यां च चिक्षेपि चण्डिकां प्रतिभूधरान् ॐ साचतां रहितास्तेन चूर्णयन्ति शिरोत्करे उवाच तं मदोद्युतमुखरागाकुलाक्षरम् ॐ देव्युवाच ॐ गर्ज गर्ज क्षणं मूढमधु यावत् पिबाम्यं मया त्वयते त्रैव गर्जिष्यन्त्याशु देवता ॐ ऋषिरुवाच ॐ एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेन कर्मकण्ठे च शूलेन मताडयत् ॐ ततः सोऽपिपदाक्रान्तस्तया निजमुखात् तदा अर्धनिष्कान्त एवासि देव्या वीरेण संवृतः ॐ अर्धनिष्कान्त एवासो युज्यमानो महासुरा तया महासिना देव्या शिरच्छित्वा निपातितः ॐ ततो हा हा कृतं सर्वं नैतदैनं नाशुत प्रहर्षं च वरं जग्मुस्तकला देवतागणाः ॐ तुष्टुस्तां सुरां देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नरुतश्चाप्तरो गणाः उत्तिश्रीमार्कण्डेयपुराणे सानुके मन्वन्तरे देवी महात्म्ये तृतीयः ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियता प्रणता स्मताम् ॐ कालाभ्राभां कटां चै अविकुलवेदां मूलिबुद्धे नुरेकां शङ्खं चक्रं कृपाणं त्रिशुकमपि करेरुद्वन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदिशपरिवृतां सेवितां सिद्धिकामैः ॐ ऋषिरुवाच ॐ शक्रादयस्तुरगणा नेतेति वीरे तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टो प्रणितं रशिरोधरां सा वाग्मिप्रहर्षबलगोत्कमजारुदेहाः ॐ देव्या यया तत्वितं जगदात्मशक्त्या निश्चेष देवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहच्च पूज्यां भक्त्या नतास्म विदतानि शुभानि सानः ॐ यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरच्च न हि वक्तुबलं बलं च सा चण्डिका किल जगत्परिपालनाय नाशाय शाशुवयस्य मतिं करोतु ॐ या श्री स्वयं सुकृतीनां भुवनेषु लक्ष्मी पापात्मनां कृतदयां हृदयेषु बुद्धिः श्रद्धा सतां कुलप्रवस्य लज्जा तां त्वा नतास्म परिपालदेवि विश्वम् ॐ किं वर्णयावतव रूपमचिन्त्य मे तत् किं चातिवीर्यमसुरक्षे गारिभूरि किं चाहवेषु चरितानि तवाति यानि सर्वेषु देवी सुरदेवगणादिकेषु ॐ हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपार सर्वाश्रयाखिलमिदं विगतं च भूतमव्याकृता हि प्रमाप्रकृतिस्त्वमाद्या ॐ यस्या समस्तसुरता समुदीरिणेन तृप्तिं प्रयासकलेषु मुखेषु देवी स्वाहा शिवै पितृणस्तु उच्चारिते त्वमतेव जनी सुधा च ॐ या मुक्तिहेतुर्विचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनीतेन्द्रे तत्त्वसारैः मोक्षातिभिर्मुनिभिरस्तसमस्तदोषैर्विद्या सा भगवते परवाहि देवी ॐ शब्दात्मिका सुनुर्जगुषा निदानम् उद्गीतरम्यपदपाठवतां च ताम्नां देवी त्रयी भगवती भोभावनाय वार्ता सर्वजगतां परमार्तिहन्त्री ॐ मेधा च देवी विदिता किल शास्त्रधारा दुर्गासु दुर्गभवसाकरसोरुसङ्गा श्रीकैटवारिहृतैककृतादिवासा गौरित्वमेव शशिमौलिकृतप्रतिष्ठा ॐ ईशस्य हासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहतमा तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण ॐ दृष्ट्वा तु देवीकृतं क्रोडीकरालं सद्यः प्राणान् ममोच महिषस्नतीव चित्रं कैर्जीवतेः कुपितान्तकदर्शनेन। ಓಂ ದೇವಿ ಪ್ರಸೀದ ಪರಮಾ ಭವತಿ ಭವಾಯ ಸದ್ಯೋ ವಿನಾಶಯ ಕೋಪವತಿ ಕುಲಾನಿ ವಿಜ್ಞಾತಮೇತದುನೈವ ಇದಸ್ತಮೇತಂ ನೀತಂ ಬಲಂ ಸುಬಿಲಂ महिषासुरस्य ಓಂ ತೇ ಸಮ್ಮತಾ ಜನಪದೇಷು ನಾಂ ತೇಷಾಂ ತೇಷಾಂ ಯಶಾಂ ಚ ಪ್ರಸೀದತಿ ಬಂಧ್ವರ್ಗः धन्यास्तैव निवृतात्मजप्रत्यधारा येषां तदापि भवति प्रसन्ना। ओं धर्म्याणि देवं सकलानि सदैव कर्माण्यत्यादृतप्रतिदिनं सुकृती करोति स्वर्गं प्रयाचितो भवति प्रसादा लोकत्रयेऽपि वरदानं देवितेन। ओं दुर्गे स्मृता हरसि भीतिमचेचयन्तो हस्ते स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका तुदन्या सर्वोपकारकरणाय सदार्धचित्ता। ओम एभिर्हतेर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेतु नूनमहितादिन्यं च देवी। ओं दृष्टैव किन्न भवति प्रकरोति भस्म सर्वासुरानर्षयत्प्रहिणोचि तत्रं लोकां प्रयान्तरिपवोऽपि क्षेत्रभूता इत्थं मतिर्भवति तेषु तेषु साध्वी। ओं खड्गप्रभानिकरविस्फुरणैतुतो ग्रेशूलाग्रकान्तिमेहिंशोऽसुराणां यन्नागतामिलेमशुमदिन्दुकण्डयोग्यानं तवै लोके तां तुदेत। ओं निवृत्तवृत्तशोनं तव देवि क्षीरं रूपं तदैतविचिन्त्यमतुल्यमन्यैः वीरं च हन्त्रः तदेव पराक्रमाणां वीरष्वकृतैव दयाते तम्। ओं केनोपमा भवत्यस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपासमरनुष्टुदाश दृष्ट्वा त्रये देवव्रदेवो नेत्रेऽपि। ओं त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीता दिवं रिपुगणाभयोऽपिवास्तम् अस्माकमन्मनिसुरारिभुवन् नमस्ते। ओं शूलेन पायिनो देवी पाहि खड्गेन चामिके घण्टासुनेन पाहि चाप्यज्वानिसुनेन च। ओं प्राच्यां रक्तप्रतीचां चण्डिके रक्षरक्षिणे ब्राह्मणेनात्मस्य उत्तरस्यां चतेश्वरी। ओं सौम्यान्यानि रूपाणि त्रैलोक्ये विचरन्ति ते यां चात्यन्तघोराणि ते रक्षात्मा तथा भुवम्। ओं खड्गशूलगदादीनि यां चात्राणि ते मिके करबलसङ्गीनि तैरस्मान् रक्ष सर्वतः। ओं ऋषिरुवाच। ओं एवं तुतासुरैर्दिव्ये कुसुमैर्नन्दनोद्भवे अर्चितां विगतां दात्रे यथा गन्धानुलेपनैः। ओं भक्त्या समत्ते त्रिदशे दिव्ये धूपे सुतोपिता प्राह प्रसादसुमके समत्तां प्रणतासुराम्। ओं देवी विवाच। ओं म्रियतां त्रिदशा सर्वे तस्मत्तोऽभिवाञ्छितम्। ओं देवावूचुः। ओं भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदेयं नियतश्चत्रुरस्माकं महिषासुरः। ओं इति चापि विरोधेयस्त्वयास्माकं महेश्वरी सन्तृता सन्तृता नो हिंसेता परमापदः। ओं यश्चमर्थस्तवीरेऽपि त्वां तोषस्त्यमलाने तस्य वित्यर्थिविभवैर्धनधारादिसम्पदाम्। ओं हृदयस्त्वत्प्रसन्ना त्वं भवेता सर्वदामिके। ओं ऋषिरुवाच। ओं इति प्रसादिता देवेर्जगतोर्थे तथात्मना तते तिक्त्वा भद्रकाली बभुवान्तरिता नृपा। ओं इत्येतत् कथितं भूपसम्भूता सायता पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। ओं पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् बुधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। ओं रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ स्वाहा। श्रीमार्कण्डेयपुराणे सार्णके मन्वन्तरे देवी माहात्म्ये चक्रादिस्तुतिर्नाम चतुर्थः। जगदम्बार्पणमस्तु। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मता। आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। दुर्गां देवीं चरणमहं प्रपद्ये। उत्तमचरितस्य रुद्रऋषेण सत्यं महासरस्वती देवता दत्तगणरूपिणी भीमाशक्ति भ्रामरी बीजं क्लीं कीलकं सूर्यस्तत्त्वं कामदमतिस्य महासरस्वती प्रदास्यते पारायणं नियोगा। ओं पादेव वाराख्येन सन्मेनार्सन्मेन अभोजामुण्डायनाकुण्ठे महेन्द्रेण पृष्ठतो ब्रह्माणेन दक्षिणविजय विष्णु वेदमवां विजय माहेश्वरेण स्कन्दयोगकुमारेण कात्यायन हृदये शिवाय न गुप्तो महाकालेन भूमौ शाकम्भरीमन्तरिक्षे कौशिके मा सर्वाङ्गे शिवाय मा स्वर्गे शमुतेजो जलज्वामानि पावक्ये महाचमुतेजो जलज्वामतोरामनाय गुरुं शाकम्भरे विकारिणे हयं भीमाय भूताय ओं रामरे ऐं क्लीं तौ अष्टवक्त्रे अष्टभुजे अष्टपादं च प्रभेदुरं चन्द्रोदं सर्वज्ञत्वत्रिमहामोहं स्वाहा। घण्टाशूलारामशङ्करं मुक्ताब्धेवचिन्दनान्तरप्रभां गौरीदेशमुपां गौरीदेशमत्तमया सा त्रिगुणाशया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणी ददौ चाशपुरेर्बाणमशले शूलचक्रवृत शङ्खघण्टे लाङ्गुलं च कार्मुकं च तराध्यायसा संविद्यापत्य सर्वज्ञत्वं प्रयच्छति। रां ह्रीं ह्रूं श्रीं क्लीं ूं चामुण्डे जयतापहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। चेतनेत्यभिधीयते। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु लज्जारूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता। नमस्तस्यै स्वाहा। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। इन्द्रियाणामधिष्ठात्रिभूतानां जागलेशया भूतेषु तं तस्यै व्याप्त्यै देवे नमो नमः। ॐ चितिरूपेण या कृस्तमेतद्व्याप्य स्थिता जगत्। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ सुतासुरैर्पूर्वमभीषसंशयत्तथासुरेन्द्रनिधिनेषु देविता करोतु सा नः शुभहेतुरेषुरेषुभानि भद्राणि विहन्तु चापदः। ॐ यासामृतं चोद्यति दैत्यतापिते यस्माभिरीचा च सुरेर्नमस्यते या च स्मृता तक्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ॐ ऋषिरुवाच स्वाहा। ॐ एवं तवाभियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यायोते ये जानव्या नृपनन्दना। ॐ सा ब्रवीतां सुरां सुभ्रभवद्भिः स्तोतेऽत्र शरीरकोशात्तास्या समुद्भूता प्रवीक्षिवा। ॐ स्तोत्रं ममैतत् क्रियते तुम्बदैत निराकृतैः देवे समेते समरे निशुम्भेन पराजितैः। ॐ शरीरकोशात्तस्या पार्वत्या निःसृतामिकां कौशिकेति समस्तेषु ततो लोकेषु गीयते। ओं तस्यां निर्गतायां कृष्णाभूतापि पार्वती कालिकेति समाख्यात हिमाचलकृताश्रया। ओं ततोमिकाम्बरं रूपं बिभ्राणां च मनोहरं ददर्शुण्डो मुण्डश्च मृत्योचुम्बनुचुम्बयो। ओं ताभ्यां चुम्भाय चाख्यात सातीव सुमनोहरा काप्याते श्रीमहाराज वासयन्ति हिमाचलम्। ओं नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां कापि सौ देवी गृह्यतां चातुरेश्वरा। ओं श्रीरत्नमतिचार्वङ्गी द्योतयन्ति तेजस्विषा सादृष्टे दैतेन्द्रां भवान् द्रष्टुमर्हति। ओं यानि रत्नानि मणयो गजाश्वादीनि मयि प्रभो त्रैलोक्ये तु समस्तानि सामृतं भान्ति ते गृहे। ओं ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजातरुष्टायां तथैवोच्चैश्रवाहयः। ओं इमानं हंससंयुक्तम् एतत्तिष्ठति दैङ्गणे रत्नभूतमिहानीतं यदासीत् वेदसोद्भुतम्। ओं निद्रे च महापद्मः समानीतो दिनेश्वरात् किञ्जल्कीनीतोचाब्धिर्मालाभं दानपङ्कजाम्। ओं चत्रन्ते वारुणङ्गेः काञ्चनत्रावितिष्ठति तथायं चन्दमरो पुरासीत् प्रजापतेः। ओं मृत्योरुक्रान्तिदानामशक्तिरे चत्वयार्ता पाशस्थलिराजस्य भ्रातुस्तव परिगृहे। ओं निशुम्भस्याब्धिजाता शतमत्ता रत्नजातया वह्निरपि ततोभ्यम् अग्निचौचे च वासति। ओं एवं दैतेन्द्ररत्नानि समत्तानि आहृतानि ते त्रैरत्नमे च कल्याणि त्वया कस्मात् न गृह्यते। ओं ऋषिरुवाच। ओं निशम्येति वचश्चुम्बस्तदा चण्डमण्डयो प्रेषयामः सुग्रीवं दूतं देव्यामहासुरम्। ओं इति एतत् वक्तव्या सा गत्वा वचनां मम यथा चाभ्येत्य सम्प्रीत्या तथा कार्यं त्वया लघुः। ओं स तत्र गत्वा यत्र ते शैलो देशेति शोभने तां च देवीं ततः प्राशक्रं मधुरया गिरा। ओं दूत उवाच। ओं देवि देतेश्वरशुम्भस्त्रैलोके परमेश्वरा दूतोऽहं प्रेषितस्येन ओं अव्याहताज्ञः सर्वासु यस्तदा देवयोनिशो निर्जिता इत्यार्षतया शृणुष्वत। ओं मम त्रैलोक्यमखिलं मम देवावशानुगा यज्ञभागानां सर्वानुपाश्नामि पृथक् पृथक्। ओं त्रैलोक्ये वररत्नानि मम वच्चान्निषेचिता तथैव गजरत्नं च हृतं देवेन्द्रवाहनम्। ओं क्षीरोदमतनोद्भूतं वच्चरत्नं ममामरे उच्चैः समसंयं तत्प्रणिपत्य समर्पितम्। ओं याञ्चान्यानि देवेषु गन्धर्वेषु उरगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने। ओं श्रीरत्नभूतां त्वां देवि लोके मन्यामहे वयं सात्वमस्मामुपागत्य रत्नोऽयम्। ओं मां वां मातुजं वापि निशुम्भं विरुविक्रमं भजत्वं चञ्चयापाङ्गि रत्नभूतासवीयतः। ओं परमेश्वरि मत्परिग्रहादेतद्बुद्ध्यात्मात्मपरिग्रहमामोद। ओं ऋषिरुवाच। ओम् इत्युक्त्वा सा तदा देवी गम्भीरान् तस्मिता जगो दुर्गा भगवती भद्रयेदं धार्यते जगत्। ओं देवी उवाच। ओं सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् योदितं त्रैलोक्याधिपतिशुम्भो निशुम्भश्चापितादृशः। ओं किं तत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धिज्वा प्रतिज्ञाया कृता पुरा। ओं यो मां जयति सङ्ग्रामे यो मे दर्पं यपोहति यो मे प्रतिपदो लोके समे भर्ता भविष्यति। ओं तदा गच्छतु शुम्भोऽत्र ओं या देवी ओं दूत उवाच। ओं नवलिप्तासंयुं तं देवी ब्रूहि कृता त्रैलोक्यमत्मातृतेन ओं अन्येषामपि दैत्यानां सर्वे देवानमीयुधे तिष्ठन्ति समुखे देवी किं पुनस्त्री त्वमेकिका। ओं इन्द्राद्या सकला देवा चतुर्येषां संयुगे शुम्भादीनां कृतं तेषां त्रिप्रिया सम्मुखम्। ओं सात्वं गच्छ मे वोक्ता पार्श्वं शुम्भनिशुम्भयो केशाकर्षणनिर्दूता गौरवामागमिष्यति। ओं देवी उवाच। ओं एवमेतद्बली शुम्भो निशुम्भश्चापि तादृशा किं करोमि प्रतिज्ञामेति नालोचिता पुरा। ओं सत्त्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृता तथा चक्त्वा सुरेन्द्राय स च युक्तं करोति यत्। श्रीमार्कण्डेयपुराणे साणुके मन्वन्तरे देवी माहात्म्ये देव्या दूतसंवादनाम पञ्चमः। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणता स्मृता। ओं नागाधिष्ठुरविष्टरां पणिपणोतं सोररत्नावलीं भासुद्वेहलतां दिवाकरनिवां नेतत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रासुचूडां परां सर्वज्ञैश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ओं ऋषिरुवाच। ओम् इत्याकरणं चौदेव्यासदूतो मर्चपूरितः समाचष्टि समागम्य दैत्यराजाय विस्तराट्। ओं तत्सदूतस्य द्वाक्यम् आकर्ण्या सुररास्तदा सक्रोधप्राह दैत्याधिपं धूम्रलोचनम्। ओं हे धूम्रलोचनाकृतं ससैन परिवारिता सामानेव दातुत्वां केशाकर्षणमतदा। ओं तत्परित्राणि दक्कश्चित् यदि ओं या देवी सर्वतव्यो मरोवापेक्षो गन्धर्व एव। ओं ऋषिरुवाच। ओं तेनाज्ञप्तः शीघ्रं तदेत्यो धूम्रलोचनावृतषष्ट्या सहस्राणां सुराणां मृतं यो। ओं सदृष्ट्वा तां ततो देवी तुहिना च तदं चिदां जगादोचे प्रियायति मूलं चुम्बनिचुम्बयो। ओं न चेत् प्रीत्यात् भवति मद्भर्तारोपेशति बलानयामि केशाकर्षणविक्कुला। ओं या देवी उवाच। ओं दैतेश्वरेण परितो बलवां बलसंवृता बलान्नसिमावेवं ततः किं ते करोम्यहम्। ओं ऋषिरुवाच। ओम् इत्युक्तस्वपिदावत्तामसुरो धूम्रलोचना ओङ्कारेणेव तं भस्मसा चकारमिका सदा। ओम् अथ क्रुद्धं महासैन्यं असुराणां तथामिका विवर्चतायिकै तीक्ष्णैः तथा शक्तिपरश्वधैः। ओं ततो दृढकोपा कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या सुवाहनः। ओम कांचित् करप्रहारिणि दैत्यानासेन चापरान् आक्रान्त चादरेणान् महासुरान्। ओम केषां चित् पाठयामासान् के कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक्। ओम छिन्नबाहुशिरतकृतास्तेन तथा परे बभूज रुद्रं कोष्ठादन्येषां पृथकेसरः। ओम क्षणे तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना। ओम श्रुत्वा नमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षेतं कृष्णं देवी केसरिणा ततः। ओम चुकोपदैत्याधिपतिशुम्भप्रस्फुरितादर आज्ञापयामास यतो चण्डमण्डो महासुरो। ओम हे चण्ड हे मुण्डबले भवे परिवारतो तत्र गच्छत गत्वा जासा समानियतां लघु। ओम केशेष्वाकृष्व बद्ध्वा वायुदिवः संशयो यदि तदा येषा विधे सर्वैरसुरैर्विनिहन्यताम्। ओम तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामतामिकाम्। उत्तिश्रीमार्कण्डेयपुराणे साणुक्ये मन्वन्तरे देवी माहात्म्ये षष्ठः। नमो देव्यै महादेव्यै शिवाय हतं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्मता। ओम ध्यायेयं रत्नपीठे शुक्लपठितं शृण्वतीं सामदाङ्गीं नस्ते काङ्घ्रिं सरोजे शशिकलधरां वल्लकीं वादयन्तीं कल्लाराबद्धमालां नियमितमिदहच्चोलिकां रक्तपत्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि बालाम्। ॐ ऋषिरुवाच स्वाहा। ॐ आज्ञप्तास्ते ततो दैत्या चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायोरभ्यद्युतायुधाः। ॐ ददृशुस्ते ततो देवीं विशद्दासामिव स्थितां सिंहस्योपलिशैलेन्द्रशृङ्गे महति काञ्चने। ॐ ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यताः कृष्टजापातिधरा ततानि तत्समीपगाः। ॐ ततः कोपं चकारोचे अम्बिका तानरेन् प्रति कोपेन चास्या वदनं श्रीवर्णो भूत्वता। ओम मृकुटीकुडला तस्य ललाटफलकादृतं कालीकरालवदनाविनिष्क्रान्तातिपाशिनी। ओम विचित्रकट्वाङ्गधरा नरमाला विभूषणा दीपचमव्रीतानुष्कुमांसातिभैरवा। ओम अतिविस्तारवलना जिह्वालनभीषणा निमग्ना रक्तनयनानादापुरितन्मुखा। ओम सा वेगेनापि वजिता घातयन्ती महासुरान् सैन्ये तत्सुरारीणामभक्षेत तद्बलम्। ओम पार्ष्णिग्राहाङ्कुशग्राहयोधघण्टा समन्वितां समादायैकहस्तेन मुखे चिक्षेपवारणाम्। ओम तथैव योधं तुरगे रतं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्तति भैरवम्। ओम एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य जैवान्यनूरसान्योपोतेत। ओम तैर्मुक्तानि शस्त्राणि महस्राणि तथा सुरैः मुखेन जग्राह रुषा दशनैर्मतितान्यपि। ओम बलिनां तद्बलं सर्वम् असुराणां दुरात्मनां ओम असिना नियता केचित् केचित् मत्वाङ्गताडिताविनाशम् असुरादन्ताग्राभेदासि। ओम क्षणे तद्बलं सर्वम् असुराणां निपातितं कालीमतिभीषणाम्। ओम शरवर्षैर्महाभीमै भीमाग्निन्ता महासुरा चादयामा चक्रैश्च मुण्डः क्षिप्तैः सहस्रजः। ओम तानि चक्राणि नैकानि विषमानानि तन्मुखं बभुर्यथार्कबिम्बानि सुबोः निगनोदरम्। ओम ततो जहासातिरुषा भीमं भैरवनादिनी काली करालवदना दुर्दर्शदशनोज्ज्वला। ओम उत्ताज महासिंहं देवी चण्डमदावता गृहीत्वा चासकेश शिरस्येनाचिनाचिनत्। ओम अतमुण्डोऽपि धावत्वां दृष्ट्वा चण्डनिपातितं तमप्यपातयात् भूमौ सा खड्गाभिहतं मृषा। ओम हतशेषं ततः सैन्यं दृष्ट्वा चण्डनिपातितं मुण्डं महावीरं दिशो भेजे भयातुरम्। ओम शिरश्चण्डच्च काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टास्तमिच्छमुभ्येति चण्डिकाम्। ओम या तावत्र चण्डमण्डो महापशो यद्यज्ञेषु शुम्भं निशुम्भं च हनिष्यसि। ओम ऋषिरुवाच स्वा। ओम तावानीतो तो दृष्ट्वा चण्डमण्डो महासुरो वाच कालीं कल्याणि चलिकं चण्डिकावचः। ओम यस्मात् चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। उत्तिश्रीमार्कण्डेयपुराणे साणुक्ये मन्वन्तरे देवी माहात्म्ये सप्तमः जगदम्बार्पणमस्तु। ओम अरुणां करुणातरङ्गाशीं शपाशां बाणस्तां मणिमादिभिरावृतां अहमित्य भावे भवानीम्। ओम ऋषिरुवाच स्वाहा। ओम चण्डे संहते दैत्ये मुण्डे च विनिपातिते बहुलेषु सैन्येषु चेतेषु सुरेश्वरः। ओम ततः कोपपराधीन चेताशुम्भप्रतापवामुद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः। ओम अद्य सर्वबलदैत्या षडशीतिरुदायुधा कम्बूनां चतुराशीति निर्यान्तु सबलैवृताः। ओं कोटिवीर्याणि पञ्चाशदुसुराणां कुलान्वेषितं कुलान् धूम्राणां निर्गच्छन्तु माज्ञया। ओं कालकादोर्द्वामोर्वा कालिकेया तथासुरा युद्धाय सज्जा निर्यान्तो आज्ञया दुरितामव। ओमित्याज्ञाप्या सुरपते शुम्भो भैरवशासना निर्जगामहस्यैन सहस्रैर्बहुभिर्वृतः। ओं आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जास्त्वने पूरयामास धरणी गगनान्तरम्। ओं ततः सिंहो महानादमतीव कृतवान् नृपा सुनेन तन्नादमम्बिका चोपब्रह्मयत्। ओं चतुर्जा सिंहघण्टानां नादापुरितन्मुखा निनादे भीषणी कालिजिज्ञे विस्तारितानाम्। ओं तं निनादोपश्रुतदैत्यैः चतुर्दिशं देवी सिंहस्तथा काली सरोजै परिवारिता। ओम् एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विता। ओं ब्रह्मेषु गुहविष्णूनां तथेन्द्रशक्तया शरीरेभ्यो विनिष्क्रम्य तद्रूपैः चण्डिकां योः। ओमस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव तच्चक्त्यसुरान्योद्यमाययो। ओं हंसयुक्तविमानाग्रे साक्षुत्रकमण्डलो आयाता ब्रह्मणे शक्तिर्ब्रह्माणि सा विधीयते। ओं माहेश्वरीवृषारूढा त्रिशूलवरधारिणी महाविलया चन्द्ररेखाय भूषणा। ओं कौमारी शक्तिस्ता च मयूरवराहना योद्धुमभ्यायो महोपिणी। ओं तथैव वैष्णवी शक्तिर्गरुडो परिसंस्थिता शङ्खचक्रगदाशाङ्गखड्गहस्ताभ्युपायो। ओं यज्ञवराहमुत्लं रूपं व्यावृतो हरे शक्तिस्थाप्यायो तत्र वाराहि बिभ्रतीं तदम्। ओं नारसिंही नरसिंहस्य बिभ्रति सदृशम् उपो प्राप्ता तत्र हटाक्षेपाक्षिप्तनक्षत्रसम्मतिः। ओं वज्रहस्ता देवेन्द्रे गजराजो परिस्थिता प्राप्ता सहस्रनयनायता चक्रस्तथैव सा। ओं ततः प्रवृतास्ताभिः देवशक्तिभिः हन्यन्तामतुरा शीघ्रं मम प्रीत्याह चण्डिकाम्। ओं ततो देवी शरीरात् विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी। ओं सा चाह धूम्रदर्शितम् ईशानोपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः। ओं ब्रूहि शुम्भं निशुम्भं च दानवामिति गर्वितो ये चान्ये दानवस्तत्र युद्धाय समुपस्थिताः। ओं त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हिर्भुजा यूयं प्रयात पातालम् इति जीवितुमिच्छता। ओं बलाबले पातति चेत् भवन्तो युद्धकाङ्क्षिणा तदा गच्छत तृप्यन्तु मच्छिवा पिशिते नमः। ओं यतो नियुक्तो दौत्येन तया देव्या शिवस्वयं शिवदूतेति लोकेऽस्मिन् ततः साख्यातिमागता। ओं तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुरा अमर्षा पूरिता जग्मुर् यत्र कात्यायिनी स्थिता। ओं ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः वर्षोद्यतामर्षां तां देवीमरारयः। ओं साजितां रहितां बाणां शूलशक्तिपरशुधां चिच्छेदिलयात्मा पुनर्मुक्तेर्महेशुभिः। ओं तस्याकृतस्तथा काली शूलपातविदारितां कट्वाङ्गभोचितां चारीन् कुर्वती विचरत्तथा। ओं कमण्डलुलाक्षेपहतवीर्यहतौजिता ब्रह्माणि चाकरो चत्रून् येनेन स्मधावति। ओं माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जकानकुमारी तथा शक्त्यातिकोपना। ओं ऐन्द्रीकुलशपातेन शतशो दैत्यदानवा पेतुर्वितरितां पृथ्व्यां रुधिरोगप्रवर्षणः। ओं तुण्डप्रहारविध्वस्ता दंष्ट्राकृत्यतवक्यता वाराहमूर्त्यानपदश्चक्रेण च विदारिता। ओं नखैर्विदारितां चान्यान् भक्षयन्ति महासुरां नारसिंही चाराजो नादापूर्णदिगम्बरा। ओं चण्डाटहासैरसुरा शिवदूत्यपितोचिता पेतु पृथिव्यां पतितां तां च गाधात सा तदा। ओं इति मातृगणं क्रुद्धं मर्दयन्तं महासुरां दृष्ट्वा पिपायैर्विविधैर्नेषु दैवारिसैनिकाः। ओं पलायनबलां दृष्ट्वा दैत्या मातृगणादितान् योद्धुमभ्याय क्रुद्धो रक्तबीजो महासुरः। ओं रक्तबिन्दुरिदा भूमौ पतत्सत्य शरीरता समुत्पतिमिन्यान् प्रवाणो महासुरः। ओं यूदेशगदापाणीन्द्रशक्त्या महासुरातश्चेन्द्रे सुवज्रेण रक्तबीजमुताडयत्। ओं क्लिशेन तस्यातु बहुश्रावणशोणितं समस्तस्तत्ततो योधा तद्रूपा तत्पराक्रमाः। ओं यावन्तः पतिताः सत्यशरीरात् रक्तबिन्दवा तावन्तः पुरुषा जाता तद्वीर्यबलविक्रमाः। ओं ते चापि यूधुस्तत्र पुरुषा रक्तसम्भवा समं मातृभितृभ्यं वज्रपातातिभीषणम्। ओं पुनश्च वज्रपातेन क्षतवस्य शिरो यदा ववाह रक्तं पुरुषा यतो जाता सहस्रजः। ओं वैष्णवे समरे चैनं चक्रेणाभिजगानः कथया ताडयामास इन्द्रितमसुरेश्वरम्। ओं वैष्णवी चक्रभिन्नस्तु रुद्रस्रावसम्भवी सहस्रचो जगद्व्याप्तुं तत्प्रमाणे महासुरैः। ओं शक्त्या जगानकौमारी वाराजितदाशना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम्। ओं स चापि गदया दैत्यः सर्वा हेवाहनत्पृथक् मात्रकोपसमाविष्टो रक्तबीजो महासुरः। ओं तस्याः तस्य बहुधा शक्तिशूलादिर्भुवे पपातयो वै रक्तौकं तेनाचं चतचोसुराः। ओं तैश्चासुराद्रक्तम्भूते असुरैः सकलं जगत् व्याप्तमासीतो देवा भयमाजग्मुरुत्तमम्। ओं तान् विषण्णां सुरां निगाप्रासत्वरं वाच कालीं चामुण्डे वित्तीर्णं मदनं कुरु। ओं मच्चत्रवाससम्भूतां रक्तबिन्दोन्महासुरां रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना। ओं भक्षयन्ति चरणे सोत्पन्नान् महासुराम् एवमे शक्षयं दैत्याक्षेण कृत्वो गमिष्यति। ओं भक्ष्यमाणः स्वया चोग्राचोत्पत्स्यन्ति चापरे इत्युक्त्वा ततो तो देवी शूलेनाभिजगानतम्। ओं मुखेन काली जगरे रक्तबीजश्च शोणितम्। ओं ततो सा वा जगानाथ कथया चतुर्चण्डिकां न चास्या वेदना चक्रे कदा पातोऽल्पिकामपि। ओं तस्याः तस्य देहात् बहु शुश्रावणशोणितं यतस्ततस्तद्वक्रेण चामुण्डा सम्प्रतीच्यते। ओं मुखे समुद्गता यस्या रक्तपातान् महासुरा तां च कादात् चामुण्डा पपौ तस्य शोणितम्। ಓಂ ದೇವಿ ಶೂಲೇನ ವಜ್ರೇಣ ಬಾಣೀರಸಭಿರಿಷ್ಟವೇ ಜಗಾನ ರಕ್ತಬೀಜಂ तं ಚಾಮುಂಡಾಪೀತಶೋಣಿತಂ. ಓಂ ಸಪಪಾತಮಹಿ ಪೃಷ್ಠೆ ಛತ್ರಸಂಗಸಮಾತಾನಿ ರಕ್ತಶ್ಚ ಮಹೀಪಾದೋ ರಕ್ತಬೀಜೋ ಮಹಾಸುರಃ. ಓಂ ತತಸ್ಯ ಹರ್ಷಮತುಲಂ ಆವಾಪತಯುಷಾನ್ ನೃಪಾ ತೇಷಾಂ ಮಾತೃಗಣೋ ಜಾತೋ ನೃತಾಶೃಂಗಮದೋದ್ಧತಃ. ಉತ್ತಿ ಶ್ರೀಮಾರ್ಕಂಡ್ಯಪುರಾಣೇ ಸಾಣುಕೆ ಮನ್ವಂತರೇ ದೇವಿ ಮಹಾತ್ಮೆ ಅಷ್ಟಮಹಾಜಗದಂಬಾರ್ಪಣಮಸ್ತು. ಓಂ ಬಂದೂಕಕಾಂಚನೇಭಂ ರುಚಿರಾಕ್ಷಮಾಲಾಂ ಪಾಶಾಂಕುಶೌ ಚ ವರದಾಂ ಚ ಬಾಹುದಂಡೈಃ ಬಿಭ್ರಾಣಮಿಂದುಶಕಲಾಭರಣಂ ತ್ರಿನೇತ್ರಂ ಅರ್ಧಾಂಬಿಕೇಶಮನಿಶಮುಪರಾಶ್ರಯಾಮಿ. ಓಂ ರಾಜೋವಾಚ. ಓಂ ಚಿತ್ರಮಿದಮಾಖ್ಯಾतं ಭಗವನ್ ಭವತಾಂ ಮಮ ದಿವ್ಯಾಶ್ಚರಿತಮಾಹಾತ್ಮ್ಯಂ ರಕ್ತಬೀಜವದಾಶ್ರಿತಂ. ಓಂ ಭೂಯೇ ಚೇಚ್ಛಾಮ್ಯಹಂ ಶ್ರೋತುಂ ರಕ್ತಬೀಜೆ ನಿಪಾದಿತೆ ಚಕಾರ ಶುಂಭೋತ್ಕರ್ಮ ಅನುಶುಂಭಶ್ಚಾತಿಗೋಪನಃ. ಓಂ ಋಷಿರುವಾಚ. ಓಂ ಚಕಾರ ಕೋಪಮತುಲಂ ರಕ್ತಬೀಜೆ ನಿಪಾದಿತೆ ಶುಂಭಾಸುರೋ ನಿಶುಂಭಶ್ಚ ಹತೆ ಶೂನ್ಯೇಷು ಚಾಹವೆ. ಓಂ ಹನ್ಯಮಾनं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यदावनिशुम्भोत मुख्यया सुरसेनया. ಓಂ ತಸ್ಯಾಗೃತಸ್ಥತಾ ಪೃಷ್ಠೆ ಪಾರ್ಶ್ವಯೋಷ್ಟಮಹಾಸುರ ಸಂದೋಷೋಷ್ಟಪುಟಾ ಕೃತ್ವಾ ಹಂತುಂ ದೇವೀಮುಪಾಯಯುಃ. ಓಂ ಆಜಗಾಮ ಮಹಾವೀರ್ಯ ಶುಂಭೋऽಪಿ ಸುಬಲೈರುತಃ ನಿಹಂತುಂ ಚಂಡಿಕಾ ಕೋಪಾತ್ ಕೃತ್ವಾ ಯುದ್ಧಂತು ಮಾತೃಭಿः. ಓಂ ತತೋ ಯುದ್ಧಮಸೀವಾಸೀತ್ ದೇವ್ಯಾ ಶುಂಭನಿಶುಂಭಯೋ ಶರವರ್ಷಮತೀವೋಗ್ರಂ ಮೇಘಯೋರಿವ ವರ್ಷತೋ. ಓಂ ಚಿಚ್ಛೇದಾಸ್ತಾತರಾಂ ತಾಭ್ಯಾಂ ಚಂಡಿಕಾ ಸುಶರೋತ್ಕರೈः ತಾಡಯಾಮಾಸಾಂಗೇಷು ಅಸ್ತ್ರೋಘೇ ಸುರೇಶ್ವರೋ. ಓಂ ನಿಶುಂಭೋ ನಿಶುತಂ ಖಡ್ಗಂ ಚರ್ಮಚಾದಾಯ ಸುಪ್ರಂ ಅದಾಡಯಂ ಮೂರ್ತಿಸಿಮಂ ದೇವ್ಯಾ ವಾಹನಮುತ್ತಮಂ. ಓಂ ತಾಡಿತೆ ವಾಹನೆ ದೇವಿ ಕ್ಷುರಪ್ರೇಣಾಸಿಮುತ್ತಮಂ ನಿಶುಂಭಸ್ಯಾಪಿ ಚಿಚ್ಚೇ ಚರ್ಮ ಚ ಪೃಷ್ಠಜನಕಂ. ಓಂ ಚಿನ್ನೇ ಚರ್ಮಣಿ ಖಡ್ಗೇ ಚಕ್ತಿಂ ಚಿಕ್ಷೇಪಸೋಸುರ ತಾಮಪ್ಯಸುಯುಧಾ ಚಕ್ರೇ ಚಕ್ರೇಣಾಯುಕಾಗತಾಂ. ಓಂ ಕೋಪಾತ್ಮಾತೋ ನಿಶುಂಭೋ ತಾಶೂಲಂ ಜಗ್ರಾಹದಾನವ ಆಯಾಂತ ಮುಷ್ಟಿಪಾತೇನ ದೇವಿ ತಚ್ಚಾಪಿ ಚೂರ್ಣಯತ್. ಓಂ ಆದಾಯತ್ಗತಾಂ ಸೋಪಿ ಷಷ್ಟಿಕಾಂ ವಿಡಿಗಾಂ ಪ್ರತಿ ಸ್ವಾಪಿ ದೇವ್ಯಾ ಶೂಲೇನ ಭಿನ್ನಾಮತ್ತುತ್ತಮಾಗತ. ಓಂ ತತಃ ಪರಶೋಸ್ತಂತಂ ಆಯಾಂತಂ ದೈತ್ಯಪುಂಗಂ ಆಹತ್ಯ ದೇವಿ ಬಾಣೌಘೈ ಅಪಾತಯತ ಭೂತಲೆ. ಓಂ ತಸ್ಮಿನ್ ನಿಪತಿತೆ ಭೂಮೋ ವಿಶುಂಭೆ ಭೀಮವಿಕ್ರಮೆ ಭ್ರಾತರೇತೀವ ಸಂಕ್ರುದ್ಧ ಪ್ರಯೋಹಂತೋಂಬಿಕಾಂ. ಸೋಂ ಸರದಸ್ತತ್ತತಾದುಚ್ಚೈ ಗೃಹೀತ ಪರಮಾಯುಧೇ ಭುಜಯುಷ್ಟಾಭಿರತಲೈ ವ್ಯಾಪ್ಯಾಶೇಷಂ ಬಭೌ ನಭಃ. ಓಂ ತಮಾಯಾಂತಂ ಸಮಾಲೋಕ್ಯ ದೇವಿ ಶಂಕಮವಾದಯತು ಜಾಶಬ್ದಂ ಚಾಪಿ ತನುತಶ್ಚಕಾರಾತೀವ ದುಸ್ಸಹಂ. ಓಂ ಪೂರಯಾಮಾಸು ಕುಭೋ ನಿಜಘಂಟಾಸುನೇನ ಚ ಸಮಸ್ತದೈತ್ಯಸೈನ್ಯಾನಾಂ ತೇಜೋಬಧವಿದಾಯಿನ. ಓಂ ತತಸ್ಸಿಂಹೋ ಮಹಾನಾದೇ ತ್ರಾಜಿತೈವ ಮಹಾಮದೇ ಪೂರಯಾಮಾಸ ಗಗಂ ಗಾಂ ತಥೈವ ದಿಶೋ ದಿಶಾ. ಓಂ ತತಃ ಕಾಲಿ ಸಮುತ್ಪತ್ಯ ಗಗಂ ಕ್ಷಾಮತಾಡಯತ್ ಕರಾಭ್ಯಾಂ ತನ್ನಿನಾದೇನ ಪ್ರಾಕ್ತುನಯಸ್ತೈ ಹಿರಾಯುಷ್ಟಾಃ. ಓಂ ಅಟ್ಟಾಟ್ಟಃ ಸಮಶಿವಂ ಶೋಧೂತಿ ಚಕಾರಃ ತೈ ಶಬ್ದೇ ಅಸುರಾತ್ರೇಷು ಶುಂಭಕೋಪಂ ಪರಂ ಯಯೋ. ಓಂ ದುರಾತ್ಮಂ ದುಷ್ಟದಿಷ್ಟೇತಿ ವ್ಯಾಜಹಾರಾಮಿಕಾಯದ ತದಾ ಜಹೇತ್ಯಭಿಹಿತಂ ದೇವಿ ಆಕಾಶತಂ ಚಿತೈಃ. ಓಂ ಶುಂಭೇನಾಗತ್ಯಜಾ ಶಕ್ತಿರ್ಮುಕ್ತ್ವಾ ಜ್ವಾಲಾತಿಭೀಷಣ ಅಯಾಂತೀವ ನಿಗೂಢಾಭಾಸಾ ನಿರಸ್ತಾ ಮಹೋಲ್ಕಯಾ. ಓಂ ಸಿಂಹನಾದೇನ ಶುಂಭಸ್ಯ ವ್ಯಾಪ್ತಂ ಲೋಕಂ ತ್ರಯಾಂತರಂ ನಿರ್ಘಾತ ಸ್ನೋ ಘೋರೋ ಜಿತವಾದಮಿನೀಪತೆ. ಓಂ ಶುಂಭಮುಕ್ತಾಂ ಚರಾಂ ದೇವಿ ಶುಂಭಸ್ತತ್ಪ್ರಹಿತಾಚರಾಂ ಚಿಚ್ಚೈಸುರೈರುಗ್ರೇಶತಜೋತತಃ. ಓಂ ತತಸ್ಸಾ ಚಂಡಿಕಾ ಕ್ರುದ್ಧಾ ಶೂಲೇನಾಬ್ಜಿಗಾನತಂ ಸದಾ ವಿಭೂತೋ ಭೂಮೋ ಮೂರ್ಛಿತೋ ನಿಪಪಾತಃ. ಓಂ ತತೋ ನಿಶುಂಭಃ ಸಂಪ್ರಾಪ್ಯ ಚೇತನಾಮಾತ್ಮಕಾರ್ಮುಕ ಆಜಗಾಮ ಶರೀರ್ದೇವೀಂ ಕಾಲೀಂ ಕೇಸರಣಂ ತಥಾ. ಓಂ ಪುನಶ್ಚ ಕೃತ್ವಾ ಬಾಹೂನಾಂ ಅಯುಧಂ ಧನುದೇಶ್ವರ ಚಕ್ರಾಯುಧೇ ನೃತ್ಯದಶ್ಚಾದಯಾಮಾಸ ಚಂಡಿಕಾಂ. ಓಂ ತತೋ ಭಗವತಿ ಕ್ರುದ್ಧಾ ದುರ್ಗಾ ದುರ್ಗಾತಿನಾಚಿನಿ ಚಿಚ್ಚೇ ದೇವಿ ಚಕ್ರಾಣಿ ಸಾಯಕಾಂ ಚ ತಾನ್. ಓಂ ತತೋ ನಿಶುಂಭೋ ವೇಗೇನ ಗದಾಮಾದಾಯ ಚಂಡಿಕಾಂ ಅಭ್ಯದಾವತ ವೈಹಂತುಂ ದೈತ್ಯಸೈನ್ಯಸಮಾವೃತಃ. ಓಂ ತಸ್ಯಾಪತತೈವಾಸು ಗದಾಂ ಚಿಚ್ಚೇ ಚಂಡಿಕಾ ಖಡ್ಗೇನ ಚಿತ್ತದಾರೇಣ ಚ ಶೂಲಂ ಸಮಾದದೆ. ಓಂ ಶೂಲಹಸ್तं समायान्तं ನಿಶುಂಭಮುರಾರ್ತनं ಹೃದಯವಿವ್ಯಾಧಶೂಲೇನ ವೇಗಾವಿದ್ಯೇನ ಚಂಡಿಕಾ. ಓಂ ಭಿನ್ನಸ್ಯ ಹೃದಯೇನ ಹೃದಯ ನಿಸ್ತೋಪರ ಮಹಾಬಲೋ ಮಹಾವೀರತಿಷ್ಠೇತಿ ಪುರುಷೋ ವದನ್. ಓಂ ತಸ್ಯ ನಿಷ್ಕಾಮತೋ ದೇವಿ ಪ್ರಹಸ್ಯ ಸನುವತ್ತತಾ ಶಿರಶ್ಚಿಚ್ಛೇದ ಖಡ್ಗೇನ ತತೋ ಸಾವತ್ವ ತದ್ಭವೆ. ಓಂ ತತಸ್ಸಿಂಹಶ್ಚಕಾದೋಗ್ರದಂ ತ್ರಾಕ್ಷುಣ್ಯ ಶಿರೋಧರಾಂ ಸುರಾಂ ತಾಂ ತಥಾ ಕಾಲೇ ಶಿವದೂತಿ ತಥಾಪರಾನ್. ಓಂ ಕೌಮಾರಿ ಶಕ್ತಿರ್ಭಿನ್ನ ಕೇಶರ್ನೇಶ್ವರ ಮಹಾಸುರ ಬ್ರಹ್ಮಾಣಿ ಮಂತ್ರಭೂತೇನ ತೋಯೇನಾನಿ ನಿರಾಕೃತ. ಓಂ ಮಾಹೇಶ್ವರಿ ತ್ರಿಶೂಲೇನ ಭಿನ್ನಾ ಪೇತುಸ್ತಥಾ ಪರೆ ವಾರಾಹಿ ತುಂಡಘಾತೇನ ಕೇಚಿಚ್ಚೂರ್ಣೀಕೃತಾ ಭವೆ. ಓಂ ಖಂಡಂ ಖಂಡಂಚ ಚಕ್ರೇಣ ವೈಷ್ಣವ್ಯಾದಾನವಾಕೃತ ವಜ್ರೇಣ ಶೈಂದ್ರಿಹಸ್ತಾಗ್ರ ವಿಮುಕ್ತೇನ ತಥಾ ಪರೆ. ಓಂ ಕೇಚಿದ್ವಿನೇಶ್ವರಸುರಾ ಕೇಚಿನ್ನಷ್ಟಾ ಮಹಾವಾದ್ ಭಕ್ತಿದಾ ಚ ಪರೆ ಕಾಲಿ ಶಿವದೂತಿ ಮೃಗಾಧಿಪೈಃ. ಉತ್ತಿ ಶ್ರೀ ಮಾರ್ಕಂಡ್ಯಪುರಾಣೇ ಸಾರ್ಣುಕೆ ಮನ್ವಂತರೇ ದೇವಿ ಮಹಾತ್ಮೆ ನವಮಹಾಜಗದಂಬಾರ್ಪಣಮಸ್ತು. ಓಂ ಉತ್ತಪ್ತೆ ಮರುಚರಾಂ ರವಿಚಂದ್ರವನ್ಯನೇತ್ರಾಂ ಧನುಶ್ಶರಯುತಾಂ ಕುಶಪಾಶುಶೂಲಂ ರಮ್ಯೈರ್ಭುಜತೀಂ ಶಿವಶಕ್ತಿರೂಪಾಂ ಕಾಮೇಶ್ವರೀಂ ಹೃತಿ ಭಜಾಮಿ ಹೃದಯದುಲೇಖಾಂ. ಓಂ ಋಷಿರುವಾಚ. ಓಂ ನಿಶುಂಭಂ ನಿಹತಂ ದೃಷ್ಟ್ವಾ ಭ್ರಾತರಂ ಪ್ರಾಣಸಂಹಿತಂ ಹನ್ಯಮಾಲಂ ಬಲಂ ಚೈವ ಶುಂಭಕ್ರುದ್ಧೋऽಭಿವೈದ್ವಚಃ. ಓಂ ಬಲಾಬಲೆ ಪಾದುಷ್ಟೇತುಂ ಮಾತುರ್ವೇಗಿರ್ಮಾನ್ಯಸಾ ಬಲಮಾಶ್ರಿತ್ಯ ಜಾತ್ಯಮಾಲಿನಿ. ಓಂ ದೇವಿವಾಚ. ಓಂ ಏಕೈವಾಹಂ ಜಗತ್ತತ್ರ ಕಾಮಮಾಪರಾ ಪಶ್ಚೈತಾ ತಟ್ಟಮಯೋಯಮಶಂತ್ಯೋ ಮದ್ವಿಭೂತಯಃ. ಓಂ ತತಃ ಸಮಸ್ತಾಸ್ತಾ ದೇವಿ ಬ್ರಹ್ಮಾಣಿ ಪ್ರಮುಖಾಲಯಂ ತಸ್ಯಾ ದೇವ್ಯಾ ತನೋ ಜಗ್ಮೋ ಏಕೈವಾಚಿತ್ತತಾಂಬಿಕಾ. ಓಂ ದೇವಿವಾಚ. ಓಂ ಅಹಂ ವಿಭೂತ್ಯಾ ಬಹುವೀರಹುರೂಪೈರದಾಚಿತಾ ತತ್ಸಂರಗಮ್ಯೇವ ತೇವಷ್ಟಿಚ್ಛಾಮ್ಯಾಚೋಸುರೋ ಭವ. ಓಂ ಋಷಿರುವಾಚ. ಓಂ ತತಃ ಪ್ರವೃತೇದ್ಯಂ ದೇವ್ಯಾ ಶುಂಭಸ್ಯ ಜೋಭಯೋ ಪಚ್ಯತಾಂ ಸರ್ವದೇವಾನಾಂ ಸುರಾಣಾಂ ಚ ದಾರುಣಂ. ಓಂ ಚರವರ್ಷೀತೈಚತ್ರೈ ತಥಾ ಚಾತ್ರೈಚು ದಾರುಣೈ ತಯೋರ್ಯದ್ನೋದ್ಭೂಯ ಸರ್ವಲೋಕಭಯಂಕರಂ. ಓಂ ದಿವ್ಯಾನ್ಯಸ್ತ್ರಾಣಿ ಸ್ವಾಮುಚೇಯಾನ್ಯತಾಮಿಕಾ ಭವಂಜತಾನ್ ದೈತ್ಯೇ ನೃಪತಿ ಘಾತಕರ್ತೃಭಿः. ಓಂ ಮುಕ್ತಾನಿ ತೇನ ಶಾಸ್ತ್ರಾಣಿ ದಿವ್ಯಾನಿ ಪರಮೇಶ್ವರೈ ಭವಂಜಲೀಲೇವೋಗ್ರಂಕಾರೋಚ್ಚಾರಣಾದಿಭಿः. ಓಂ ತತಃ ಶರಹತೈರ್ದೇವಿ ಮಾಚ್ಛಾದಯಿತಸೋಸುರಾ ಸಾಪಿ ತತ್ಪಿತಾ ದೇವಿ ಧನುಶ್ಚಿಚ್ಛೇದಚಿಚ್ಭಿः. ಓಂ ಚಿಹ್ನೆ ಧ್ವಂಸಜೈತೇಂದ್ರ ಶಕ್ತಿಮತಾ ತದೇ ಚಿಚ್ಚೇ ದೇವಿ ಚಕ್ರೇಣ ಸ್ಥಿತಾಂ. ಓಂ ತತಃ ಖಡ್ಗमुपादाय ಶತೇಂದ್ರಂ ಚ ಭಾನುಮತ್ ಅಭ್ಯಧಾವತತಾಂ ದೇವೀಂ ದೈತ್ಯಾನಾಂ ಅಧಿಪೇಶ್ವರಃ. ಓಂ ತಸ್ಯಾಪತತೈವಾಸು ಖಡ್ಗಂ ಚಿಚ್ಚೇದ ಚಂಡಿಕಾ ಧನುರ್ಮುಕ್ತೆ ಹಿತೈರ್ಬಾಣೈ ಚರ್ಮಶಾರ್ಕಕರಾಮಲಂ. ಓಂ ಅಶ್ವಾಂ ಚ ಪಾತಯಾಮಾಸ ರಥಂ ಸಾರಥಿನಾ ಸಹ ತಾಶ್ವಸತಾ ದೈತ್ಯಾ ಛಿನ್ನದನ್ವಾಂ ಸಾರಥಿಃ. ಓಂ ಚಗ್ರಾಮುದ್ಗರಂ ಘೋರಂ ಅಂಬಿಕಾ ನಿರ್ನೋದ್ಯತಾ ಚಿಚ್ಚೇದಾಪತತಸ್ಯ ಮುದ್ಗರಂ ನಿಶಿತೈಶರೈಃ. ಓಂ ತಥಾಪಿ ಸ್ವಪಿತಾವತ್ತಾಂ ಮುಷ್ಟಿमुद्यम्य वेगवान् समुष्टिं पादयामास हृदये दैत्यपुङ्गवः. ಓಂ ದೇವ್ಯಾಸ್तं चापि सा देवी तनेनोरस्य ताडयतो ततः प्रहारापि हतो निपपातमहीतले. ಓಂ ಸದೈತ್ಯರಾಜ ಸಹಸಾ ಪುನರೇವ ತತೋತ್ಥಿತಾ ಉತ್ಪತ್ತಿ ಚ ಬೃಹದ್ಯೋಚಿದೇವೀಂ ಗಗನಮಾಸ್ಥಿತಃ. ಓಂ ತತ್ರಾಪಿ ಸಾ ನಿರಾಧಾರಾಯುಧೇ ತೇನ ಚಂಡಿಕಾ. ಓಂ ನ್ಯುದ್ಧಂಕೆ ತಥಾ ದೈತ್ಯಶ್ಚಂಡಿಕಾ ಚ ಪರಸ್ಪರಂ ಚಕೃತಪ್ರತಿಮಂ ಸಿದ್ಧಿಮುನಿವಿಸ್ಮಯಕಾರಕಂ. ಓಂ ತತೋ ನಿತುಂದಂ उत्पाट्य भ्रामयामास शिक्षेप धरणीतले. ओं सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यधावत दुष्टात्मा चण्डिके तनुनेच्छया. ओं तमायान्तं ततो देवी सर्वदैत्यनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि. ओं सगता सोपादौर्यां देवी शूलाग्रविख्यता चालयं सकलां पृथ्वीं साप्तिदीपां च पर्वताम्. ओं ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मने जगत्स्वास्थ्यमतीवाप निर्बलं चाभवन्नभः. ओं उत्पातमेका शोल्काये प्राकाशं तेषमं यो सरितो मार्गवाहिन्यस्तथा त्वं तत्र पातते. ओं ततो देवगणाः सर्वे हर्षनिर्भरमानसा बभूर्निहते तस्मिन् गन्धर्वायितं जगुः. ओं आवादयं तथैवान्ये नृतुश्चाप्तरो गणा ओं पुण्यस्तथा वाता सुप्रभो भूद्दिवाकरः. उत्तिश्रीमार्कण्डेयपुराणे सानुक्यमन्वन्तरे देवी माहात्म्ये दशमः जगदम्बार्पणमस्तु. सत्याः सन्तु यजमानस्य कामाः. वाद्यम्. ओं बालरविद्युतबिन्दुकिरीटां तुङ्गकुचां नयनत्रतयुक्तां स्मैरमुखीं वरदां कुचपाशां भीतिकरां प्रभजे भुवनेशीम्. ಬರಡೆ ಎಂಚಲ. ऋषिरुवाच स्वाहा. ॐ देव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरावन्यपुरोगमात्ता कात्यायनीं तुष्टुवृक्षलाभाविकासितप्राज्यविकासिता च. ॐ देवी प्रपन्ना तेरे प्रसीदा प्रसीदमातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं तुमेश्वरी देवी चराचरस्य आधारभूता जगदत्वमेका महीस्वरूपेण इतस्थितासि. अपां स्वरूपस्तया दये दत्ताभ्यासे कृष्णमलङ्घ्यवीर्ये. ॐ त्वं वैष्णवी शक्तिरन्तवीर्या विच्युच्च बीजं परमात्माया सम्मोहितं देवि समस्तमे तत्त्वं वै प्रसन्ना वै मुक्तिहेतुः. त्वमिद्या समस्ता सकला जगत्सु एकया पूरितं वै दत्ता ते तिष्ठव परापरोक्तिः. सर्वभूताय दादे मुक्तिमुक्तिप्रदायिने त्वं तु एका वा भवन्तु परमोक्तयः. सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तु ते. ॐ कलाकाष्ठादिरूपेण परिणामप्रदायिने उच्चत्य वरदो शक्ते नारायणि नमोऽस्तु ते. ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते. ॐ सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तु ते. ॐ शरणागतदीनार्थपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तु ते. ॐ हंसयुक्तयुमानस्ते ब्रह्माणि रूपधारिणि कौशाम्बहच्चरिके देवी नारायणि नमोऽस्तु ते. ॐ त्रिशूलचन्द्रायुधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तु ते. ॐ मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंताने नारायणि नमोऽस्तु ते. ॐ शङ्खचक्रगदाचार्गगृहीतपरमायुधे प्रसीदवैष्णवी रूपे नारायणि नमोऽस्तु ते. ॐ गृहीतोऽग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्दरे वरारूपिणि शिवे नारायणि नमोऽस्तु ते. ॐ नरसिंहरूपेणोग्रेण हन्तं दैत्यां कृतोद्यमे त्रैलोक्यत्याणसहिते नारायणि नमोऽस्तु ते. ओं किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चेन्द्रे नारायणि नमोऽस्तुते। ओं शुभदूती स्वरूपेण हतिदैत्य महाबले घोररूपे महामरावे नारायणि नमोऽस्तुते। ओं दंष्ट्राकरालवदने चिरोमाला विभूषणे चामुण्डे मुण्डमतने नारायणि नमोऽस्तुते। ओं लक्ष्मीलज्जे महाविद्ये चध्ये पट्टिसुते ध्रुवे महारात्रि महामाये नारायणि नमोऽस्तुते। ओं एते सरस्वतिवरे भूतिवाभ्रमितामसि एते त्वं प्रसीदे चै नारायणि नमोऽस्तुते। ओं सर्वत्वरूपे सर्वे चै सर्वशक्तिसमन्विते भयमित्रायिनो देवि दुर्गे देवि नमोऽस्तुते। ओं एतत्ते भुजनं सौम्यं लोचनत्रयभूषितं पाचनः सर्वभूतेभ्यः कात्यायनि नमोऽस्तुते। ओं ज्वालाकरालमत्युग्रमचेजासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते। ओं हिनस्थिदैत्यतेजां जुसुनीना पूरया जगत् सा गण्डा पातु नो देवी पापेभ्यो न सुतानिव। असुरासृग्वसा पङ्कचर्चितस्येकरोज्ज्वलः बाह्यखड्गो भूतु चण्डिके त्वानुता वयम्। ओं रोगानचेचा न पतन्ति तुट्टारुट्टादुकामां सकलानभीष्टान् त्वामाचितानानविपन्नराणां त्वामाचितां ह्याश्रयतां प्रयान्ति। ओं एतत्कृतं यत्कथनं तयाद्या धर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वामिके तत्प्रकरोति कान्या। त्वां विद्याशास्त्रेषु विवेकदीपेष्वाद्ये च वाक्येषु च घातुधन्या ममत्वकृत्येति महान्धकारे ब्राह्मयस्येतोतीव विश्वम्। ओं रक्षांसि यत्रोग्रविचाचनागा यत्रारयोदस्ति बलानि यत्र दावानलो यत्र शताब्दिमध्ये तत्र स्थिता त्वं परिभाति विश्वम्। ओं विश्वेश्वरी त्वं परिभाति विश्वं विश्वात्मिका धारयसि इह विश्वं विश्वेच्च वन्द्या भवती भवन्ते विश्वात्रयामे त्वयि शक्तिनम्रा। ओं देवि प्रसीद परिपालय नोरिवीते नित्यं यथा सुरवदातु नैव सद्यः पापानि सर्वजगतां प्रशमं नयाचोत्पादपाकमितां च महोपसर्गान्। ओं प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणे त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव। ओं देवी वाच। ओं वरदां दुर्गणां रम्यं हंसेच्युता त्वं ऋणध्वं प्रयच्छां जगतामुपकारकम्। ओं देवा ऊचुः। ओं सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमत्मद्वैर्विनाशितम्। ओं देवी वाच। ओं वैवस्वतेन्द्रे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्यानुत्पत्स्येते महासुरो। ओं नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्थो नाच इच्छामि विन्ध्याचलनिवासिनी। ओं पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि विपरीतां च दानवान्। ओं भक्षयत्याचतानुग्राम विप्रयुक्तान् महासुरान् रक्तादन्तापि विच्छन्ति दाडिमी कुसुमोपमा। ओं ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्यारिष्यन्ति सोतं रक्तदन्तिकाम्। ओं भूयश्च वार्षिक्यमनावृष्ट्यामनम्बति मुनिभिः संसृता भूमौ सम्भविष्यामि योनिजा। ओं ततश्शतेन नेत्राणां निरीक्षिष्याम्यहं मुनिं कीर्तयिष्यन्ति मनुजाक्षताक्षीमिति मां तथा। ओं ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराशाकैरावृष्टे प्राणधारकैः। ओं शाकम्भरीति विख्यात्मता यास्याम्यहं भुवि। ओं तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवेति विख्यातं तन्मे नाम भविष्यति। ओं पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि वक्तयिष्यामि मुनीनां त्राणकारणात्। ओं तदा मां मुनयः सर्वे तोचन्त्या नम्रमूर्तयः भीमादेवेति विख्यातं तन्मे नाम भविष्यति। ओं यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं ब्राह्मणं रूपं कृत्वा शङ्केय षट्पदम्। ओं त्रैलोक्यस्यैतार्थाय वदिष्यामि महासुरं ब्राह्मरीच मां लोका तदा तोचन्ति सर्वदा। ओं इत्थं यदा यदा बाधा दानवत्ता भविष्यति तदा तदावतीर्याहं करिष्याम्यरिसंशयम्। त्वत्तिश्रीमार्कण्डेय पुराणे सार्णिके मन्वन्तरे देवी माहात्म्ये नारायणस्तुतिर्नाम एकादशः। जगदम्बार्पणमस्तु। ओं विद्युद्धां समप्रभां भगवती स्कन्दस्थितां भीषणां कन्याभिकरवालकेटविलसद्दस्ताभिरासेवितां हस्ते चक्रगदासि केटविशिखां चापं गुणं तर्जनीं बिभ्राणां नीलात्मिकां श्रीधरां दुर्गां त्रिनेत्रां भजे। ओं देव्युवाच। ओं एभिस्तवैष मां नित्यं तोचते समाहितः तस्यां सकलां बाधां शमयिष्यामि संशयम्। ओं मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति तद्वद्वदं शुम्भनिशुम्भयोः। ओं अष्टम्यां चतुर्दश्यां नवम्यां चैकचेतसः शोषन्ति चैवे भक्त्या मम माहात्म्यमुत्तमम्। ओं न तेषां दुष्कृतं किञ्चित् दुष्कृतोऽथ न चापतः भविष्यति न दारिद्र्यं चैवेष्टवियोजनम्। ओं शत्रुभ्यो न भयं तस्य तस्थितो वा न राजतः न शत्रा न दोयोगात् कदाचित् सम्भविष्यति। ओं तस्मा ममेतं माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च भक्त्या परं स्वत्तयनं महत्। उपसर्गानशेषां तु महामारी समुद्भवां तदा त्रिविधमुत्पातं माहात्म्यं शमयन्व। ओं यत्रे तत्पठ्यते सम्यक् नित्यमाय तदनेम वा सदा नित्यं भोक्ष्यामि सान्निध्यं तत्र मे स्थितिम्। ओं बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं मयितं महात्म्यमुच्चार्यं श्राव्यमेव च। ओं जानता जानता वापि बलिपूजामिता कृतां प्रतिशिक्षाम्यं प्रीत्या वह्निहोमं तथा कृतम्। ओं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां मयितं महात्म्यं श्रुत्वा भक्तिसमन्वितः। ओं सर्वबाधाविनिर्मुक्तो धनधान्यसुतान्विता मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ओं श्रुत्वा ममीतं महात्म्यं तथा चोत्पत्तयश्च पराक्रमं च विद्येषु जायते निर्भयः पुमान्। ओं रिपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं शृण्वताम्। ओं शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने गृहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम। ओं उपसर्गासु मम्यां च गृहपीडा च दारुणा दुःस्वप्नं च निर्वदृष्टं दुःस्वप्नमुपजायते। ओं बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे नृणां मैत्रीकरणमुत्तमम्। ओं दुर्वृत्तानां शेषाणां बलहानिकरं रं रक्षोभूतपिशाचानां पठना देवनाशनम्। ओं सर्वं ममैतं माहात्म्यं मम सन्निधिकारकम्। ओं पशुपुष्पार्घधूपैश्च गन्धदीपैः ततोत्तमैः प्राणां भोजनैः होमैः प्रोक्षणैरहर्निशम्। ओं अन्ये च विधे भोगे प्रदाने वत्सरेण या प्रीतिर्मे कृते सास्मिन् सकृद्दुच्चरितेषु ते। ओं श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम। ओं विद्येषु धृतं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् त्वदेवैर्कृतं वैपुंसा न जायते। ओं युष्माभिस्तयतो याश्च ब्रह्मर्षिभिः ब्रह्मणादिकृता ता तु प्रयच्छन्तु शुभां मतिम्। ओं अरण्ये प्रान्तरे वापि दावाग्निपरिवारिता दस्युभिर्वावृतशून्यो गृहीतो वापि शत्रुभिः। ओं सिंहव्याघ्रानुयातो वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्जप्तो बध्योबन्धगतोऽपि वा। ओं आगूर्णितो वा वातेन सतपोते महार्णवे पतत्वजापि शत्रेषु सङ्ग्रामे वृषदारुणे। ओं सर्वबाधासु घोरासु वेदनाभ्यर्थितो भवा स्मरं ममैतच्चरितं नरो मुच्यैत सङ्कटात्। ओं मम प्रभावसिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरितश्चरितं मम। ओं ऋषिरुवाच। ओम् इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत। ओं तेऽपि देवा निरातङ्का स्वाधिकाराधिता पुरा यज्ञभागपुरश्चर्वे चक्रुर्विनिहतारयः। ओं दैत्या च देव्या निहते शुम्भे देवीरुपयुजे जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे। ओं निशुम्भे च महावीरे शेषा पातालमायुः। ओं एवं भगवती देवी सा नित्या विपुनः पुनः सम्भूय कृते भूपजगतः परिपालनम्। ओं त्वये तन्मोयते विश्वं तैव विश्वं प्रसूयते सा याचिदात विज्ञां तुष्टारद्यं प्रेच्छति। ओं व्याप्तं ते तत्सकलं ब्रह्माण्डं अनुजेश्वरा महादेव्या महाकाली महामारी स्वरूपया। ओं शैव काले महामारी सव्यसृष्टिर्भवत्यदा स्थितिं करोति भूतानां शैव काले सनातनी। ओं भवकाले नृणां शैवा लक्ष्मीवृद्धिप्रदा गृहे शैवा भावे तथा लक्ष्मीर्विनाशायोपजायते। ओं स्तुता सम्पूजिता पुष्पै गन्धधूपादिभिस्तथा ददाति वित्तं पुत्रां च मतिं धर्मे गतिं शुभां। सत्यश्रीमार्कण्डेयपुराणे सार्णिके मन्वन्तरे देवी माहात्म्ये भगवती वाक्यं नाम द्वादशः जगदम्बार्पणमस्तु। ओं बालार्कमण्डलाभासां चतुर्बाहं त्रिलोचनां पाशाङ्कुचराभीतिं धारयन्तीं शिवां भजे। ओं ऋषिरुवाच स्वाहा। ओं एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम्। ओं एवं प्रभावा सा देवेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमाया। ओं त्वया तु मेष वैश्चैतथैवान्ये विवेकिनः मोक्यन्ते मोहिताश्चैव मोहमेशन्ति चापरे। ओं तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता शैव नृणां भोगस्वर्गापवर्गदा। ओं मार्कण्डेय उवाच। ओं इति तत्तवचः श्रुत्वा सुरतः सनराधिपः प्रणिपत्य महाभागं संश्रितं च व्रतव्रतम्। ओं निरुण्णोति ममत्येन राज्यापहरणेन च जगामसद्यस्तपते च वैशो महामुने। ओं सन्दर्शनार्थमम्बाय निधिपुलितमास्थितः स च वैशस्तपत्ते पे देवी सूक्तं परं जपन्। ओं तौ तस्मिन् बलिने देवे कृत्वा मूर्तिं महीमहीमर्हणां चक्रदूतस्या पुष्पधूपाग्नितर्पणैः। ओं निराहारोहितात्मानो तन्मनस्कौ समाहितो दूतस्थो बलिं चैव गात्रातृकुक्षितम्। ओं एवं समाराधयतो स्त्रीभिर्वैश्यैर्यतात्मनो परितुष्टा जगद्धात्री प्रत्यक्षं प्राहचण्डिका। ओं देव्युवाच। ओं यत्प्रार्थते त्वया भूपा त्वया जगदनन्दनामत्तत्प्राप्यतां सर्वं परितुष्टा ददामि ते। ओं मार्कण्डेय उवाच। ओं ततो व्रे नृपो राज्यमिभ्रंशन्यजन्मनि अत्रैव च राज्यं हतिशत्रुबलं बलात्। ओं सोऽपि वैशस्ततो ज्ञानं बव्रे निर्विण्णमानसः ममेत्यमिहिति प्राज्ञसङ्गविच्युतिकारकम्। ओं देव्युवाच। ओं स्वल्पैरहोभिर्नृपते सम्राज्यं प्राप्स्यते भवान्। ओं हत्वा रिपूनस्खलितं तव तत्र भविष्यति। ओं मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः। ओं सावर्णिको मनुर्नाम भवान् भुवि भविष्यति। ओं वैश्यवर्यत्वया यश्च वरत्नत्वोऽभिवाञ्छितः। ओं तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। ओं मार्कण्डेय उवाच। ओमिति दत्त्वा तयोर्देवी यदा विलशतं वरं बभुवान्तरस्ता सद्यो भक्त्या ताभ्यामभिट्टुता। ॐ एवं देव्या वरं लब्ध्वा सुरतक्षत्रियर्षभः सूर्याजन्मसमासाद्य सावरणिर्भविता मनुः। ॐ इति दत्त्वा तयोर्देवी यदा विलसितं वरं बभुवान्तरयिता सद्यो भक्त्या ताभ्यामभिट्टुता। ॐ एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभः सूर्याजन्मसमासाद्य सावर्णिर्भविता मनुः। क्लीं ॐ स्वाहा महासरस्वत्याय नमः। श्रीमार्कण्डे पुराणे सार्णिके मन्वन्त्रे देवी महात्मे सुरतवैश्ययोर्प्रदातं नाम त्रयोदशः। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पता। ॐ वैश्वोऽपि सर्वसङ्गेभ्यो निर्वृत्तो ज्ञानमातितः रागाद्दोषनिर्मुक्ता पुनर्योगमपैवान् इति सुरतनरेन्द्रभक्तियोगं कथयति यश्च शृणोति भक्तियुक्तः युमलमतिरुपास्य योगवेगं मुदितमनादिविजैः मोदतेषु समाधिवैशेन्द्र समाधियोगं समाधियुक्तः सतं शृणोति यः समाधिभङ्गं भवेत् समाधियां सिद्धिर्भवतु मे देवी तत्प्रसादान्नेश्वरी सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। ॐ अहं रुद्रेभिर्वसो विस्तराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भाविभिर्महमिन्द्राग्नि अहमच्युनोभा अहं सोमामाहसं बिभर्म्यहं चत्वारमुतभूषणं भगम् अहं दादामित्रवीणम् अभित्पाते सुप्राव्ये यजामानाय सुन्वते अहं राष्ट्रे सङ्गमाने वसोनां चतुर्दशे प्रथमा यज्ञानां तां मा देवाव्यदधपुरत्र भूरिस्तात्रां भूर्या वेचयन्ति मया सो अन्नामज्ञो उपस्याति यप्राणीति यैं शृणोत्युक्तम् अमन्तवो मां तव पक्षियन्त्यच्युदिच्चो तच्चद्दिवन्ते वदामि अहमेव त्वयमिदं वदामि जिष्टं देवेभिरुतमानुषेभिः यं कामयेतं तामग्रं कृणोमि तं ब्रह्माणं तमृषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विजेशरावे हन्तवाहु अहं जनाय समसं कृणाम्यहं द्यावाः पृथिवी आविवेश अहं दुवे पितरानस्य। ब्रह्मणोपस्पृशामि। अहमेव वाचा इव प्रवाम्यारभामाणा भुवानानि विश्वा परो दिवा परयेन पृथिव्यै तावती महिना सम्बभूव। ॐ हिरण्यवर्णां हरिणीं सुवर्णरथस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं देयङ्गम् पूर्वामृतमद्याम् अस्तिनादप्रमोदिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी द्विषतां तां तस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं प्रपद्ये तां त्वां आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च भाग्या लक्ष्मीः उपैतु मां देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। कृत्तिवासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्णुत मे गृहात्। गन्धद्वारां दुरादर्शामुष्टपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं मनसक्काममाकोतिं वाचः सत्यमसीमहे। पशूनां रूपमन्नस्य मैत्रीतां सह कर्दमेन प्रजा भूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपत्सृजन्तु स्निग्धानि चिक्लीतव समे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं सुवर्णामेव मालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः। आर्द्रां यत्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। तां महावह जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। यस्य च प्रयतो भूत्वा जुहुयादाज्यमन्महं श्रियपञ्चजहर्षञ्च श्रीकामस्य ततं जपेत्। त्वदायी गोदायी धनधायी महाधने धनं मे दिशतां देवी सर्वकामां च देहि मे। पुत्रपौत्रधनं धान्यं मत्स्यश्वादिगवेरतम् प्रजानां भवसि माता आयुष्मन्तं करोतु मां। न क्रोधो न समाश्चर्यं न लोभो न सुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्। चन्द्राभां लक्ष्मीमीचानां सूर्याभां श्रियमैश्वरीं चन्द्रसूर्याग्निवर्णाभां श्रीमहालक्ष्मीमुपास्महे। धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते। वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनाः। वर्षन्तु ते विभावरि दिवो अभ्रस्य विद्युताः। रोहन्तु सर्वबीजान्यवब्रह्मद्युषो जहि। पद्मानने पद्मौरु पद्माक्षी पद्मसंभवे। तन्न भजत्वपद्माच्चेन सौख्यं लभाम्यहम्। पद्मप्रिये पद्मिनि पद्मास्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व। महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। सरसिजनिलये सरोजहस्ते धवलतरां भगवति हरिवल्लभे त्रिभुवनभूतिकरे प्रसीदमख्यं या सा पद्मासनस्था विपुलघटितरे सद्यवत्रायताक्षी गम्भीरा वर्तनाभिस्तनवरनमिता सुप्रवस्तोत्तरीया नित्यं सा पद्महस्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायण नमोऽस्तुते। ॐ। अथ कल्पोक्तपूजां करिष्ये। ॐ दुर्गां भगवतीं ध्यायेत् मूलमन्त्रादिदेवतां वाणीं लक्ष्मीं उमां देवीं महामायां विचिन्तये महिषग्नीं दशभुजां कौमारीं सिंहवाहिनीं दानवां तर्जयन्ते च सर्वकामदुगां च वा। श्रीदुर्गायै नमः। ध्यायामि ध्यानं समर्पयामि। वाक्त्रिदुर्गादिरूपेण विश्वमावृत्वतिष्ठसि आवाहयामि त्वां देवी सम्यक् सन्निहिता भव। श्रीदुर्गायै नमः। आवाहनं समर्पयामि। भद्रकाली नमस्तेऽस्तु भक्तानां ईप्सितार्थते स्वर्णसिंहासनं चारुप्रीत्यर्थं प्रतिगृह्यतां। श्रीदुर्गायै नमः। आसनं समर्पयामि। सर्वस्वरूपे सर्वे सर्वशक्तिसमन्विते कृताञ्जलिपुटो भक्त्या स्वागतं कल्पयाम्यहं। श्रीदुर्गायै नमः। स्वागतं समर्पयामि। महालक्ष्मी महामाये महाविद्यास्वरूपिणी अर्घ्यपाद्याचनां देवी गृहाण परमेश्वरी। श्रीदुर्गायै नमः। अर्घ्यपाद्य आचमनानि समर्पयामि। दूर्वाङ्कुरसमायुक्तं गन्धादिसुमनोहरं मधुवर्कं मया दत्तं नारायणि नमोऽस्तुते। श्रीदुर्गायै नमः। मधुवर्कं समर्पयामि। स्नानं पञ्चामृतं देवी भद्रकाली जगन्मयी भक्त्या निवेदितं तुभ्यं विश्वेश्वरि नमोऽस्तुते। श्रीदुर्गायै नमः। पञ्चामृतस्नानं समर्पयामि। आप्यायस्तु तमे सुते विच्युतत्ववृष्टिं भवावाजत्यसङ्गते तदिक्राव्णो अकारिजं जुष्टारक्षत्यवाजिनः सुरभिनोमुखाकरत्प्रणायों चिदार्हत। घृतं मीमिक्षे घृतमत्ययो निर्घृते चितो घृतं मुच्यधाम अनुच्यतमावाहमादयत्य स्वाहा। घृतं मृगवक्ति हव्यं मधुवातारतायते मधुक्षरन्ति सिन्धावः माद्यैर्नश्चन्तो च धीः। स्वादुप्पावत्वदिव्याय जन्माने स्वादुरिन्द्राय सुहवेतु नाम्ने स्वादुरमित्राय वरुणाय वायवे बृहस्पताय मधुमानदाभ्यः। याप्पलिनीर्याफला विश्वायाश्च विष्णुनेः बृहस्पतिप्रदूतास्तानो मञ्चन्तं मासः। शुद्धोदकसमायुक्तं गङ्गासलिलमुत्तमं स्नानं ग्रहाण देवेश भद्रकाय नमोऽस्ते दुर्गाय मा शुद्धोदकस्नानं समर्पयामि। वस्त्रं ग्रहाण देवेश देवाङ्गसदृशं नवं विश्वेश्वरि महामाये नारायणि नमोऽस्तुते। श्रीदुर्गायै नमः। वस्त्रयुग्मं समर्पयामि। गोदावरी नमस्तुभ्यं सर्वाभीष्टप्रदायिनि सर्वलक्षणसम्भूते दुर्गादेवी नमोऽस्तुते। श्रीदुर्गायै नमः। कञ्चुकं समर्पयामि। तक्षकादन्तकर्कोटनागयज्ञोपवीतिनि सवर्णं यज्ञसूत्रं तीर्थानि हरिवासिनि। श्रीदुर्गायै नमः। स्वर्णयज्ञोपवीतं समर्पयामि। नानारत्नविचित्राढ्यां मलयां सुमनोहराम् अलङ्कारां ग्रहाणत्वं ममाभीष्टप्रदा भव। श्रीदुर्गायै नमः। आभरणानि समर्पयामि। गन्धं चन्दनसंयुक्तं कुङ्कुमादिमिश्रितं ग्रहाणदेवी लोकेषु जगन्मातृ नमोऽस्तुते। श्रीदुर्गायै नमः। गन्धं समर्पयामि। बिल्ववृक्षकृतावासे बिल्वपत्रप्रिये शुभे बिल्ववृक्षसमुद्भूते गन्धस्य प्रतिरक्षतां। श्रीदुर्गायै नमः। बिल्वगन्धं समर्पयामि। अक्षतां विपदां देवहरिद्राचूर्णमुखितां। गणेशकं दुर्गा अक्षतां समर्पयामि। मालती बिल्नुन्दार कुन्दजाते मिश्रितं पुष्पं ग्रहाण देवेश सर्वमङ्गलदा भव। शिवपत्नी शिवे देवी शिवभक्तभयापहे द्रोणपुष्पं मया दत्तं ग्रहाण शिवदा भव। श्रीदुर्गाय नमः। पुष्पाणि समर्पयामि। ॐ वाराख्यै नमः। पादौ अङ्गपूजां करिष्ये। ॐ वाराख्यै नमः। पादौ पूजयामि। ॐ चामुण्डायै नमः। जङ्घे पूजयामि। ॐ माहेन्द्राय नमः। जानुनी पूजयामि। ॐ वागीश्वर्यै नमः। उरु पूजयामि। ॐ ब्राह्मे नमः। गुह्यं पूजयामि। ॐ कालरात्र्यै नमः। कटिं पूजयामि। ॐ जगन्मायाय नमः। नाभिं पूजयामि। ॐ माहेश्वर्यै नमः। कुक्षिं पूजयामि। सरस्वती नमः। हृदयं पूजयामि। कात्यायनी नमः। कण्ठं पूजयामि। शिवदूते नमः। हस्तान् पूजयामि। नारदिम्मे नमः। बाहुं पूजयामि। इन्द्राणीं महामुखं पूजयामि। शिवाय नमः। नासिकां पूजयामि। यथाक्षे नमः। कर्णौ पूजयामि। त्रिपुरहन्त्रे नमः। नेत्रत्रयं पूजयामि। परमेश्वरे नमः। ललाटं पूजयामि। शाकम्भरे नमः। शिरः पूजयामि। कौशिक्ये नमः। सर्वाणि अङ्गानि पूजयामि। श्रीवृक्षोद्भूतं महादेवी प्रियं सुधा बिल्वपत्रं प्रयच्छामि। पवित्रं सुरेश्वरी दुर्गाय नमः। बिल्वपत्रं समर्पयामि। पुष्पपूजां करिष्ये। ॐ दुर्गाय नमः। तुलसीपुष्पं समर्पयामि। कात्यायनी नमः। चम्पकपुष्पं समर्पयामि। कौमारी नमः। जातिपुष्पं समर्पयामि। काली नमः। केतकीपुष्पं समर्पयामि। गौरी नमः। करवीरपुष्पं समर्पयामि। लक्ष्मी नमः। उत्पलपुष्पं समर्पयामि। सर्वमङ्गलाय नमः। मल्लिकापुष्पं समर्पयेन्द्राणि ऋतुकापुष्पं सरस्वती श्रीभगवते सर्वाणि पुष्पाणि समर्पयामि। चतुष्षष्टियोगिनि पूजां करिष्ये। ॐ जयायै नमः। ॐ विजयायै नमः। ॐ जयन्ते नमः। ॐ अपराजितायै नमः। ॐ दिव्ययोगिन्यै नमः। ॐ सिद्धयोगिन्यै नमः। ॐ महायोगिन्यै नमः। ॐ गणेश्वर्यै नमः। ॐ प्रेतवासिन्यै नमः। ॐ डाकिन्यै नमः। ॐ शाकिन्यै नमः। ॐ कालिक्यै नमः। ॐ कालरात्र्यै नमः। ॐ निशाचर्यै नमः। ॐ वेताल्यै नमः। ॐ रौद्रकाल्यै नमः। ॐ भुवनेश्वर्यै नमः। ॐ ऊर्ध्वकेश्यै नमः। ॐ विरूपाक्ष्यै नमः। ॐ कूष्माण्ड्यै नमः। ॐ नरभोजिन्यै नमः। ॐ वटकायै नमः। ॐ वीरभद्रायै नमः। ॐ राक्षस्यै नमः। ॐ कलहप्रियायै नमः। ॐ धूम्राक्ष्यै नमः। ॐ घोररक्ताक्ष्यै नमः। ॐ विश्वरूपायै नमः। ॐ भयङ्कर्यै नमः। ॐ वीरकौमार्यै नमः। ॐ चण्डायै नमः। ॐ वाराख्यै नमः। ॐ मुण्डधारिण्यै नमः। ॐ ध्वंसिन्यै नमः। ॐ मुख्यै नमः। ॐ धूम्राण्यै नमः। ॐ प्रेतवासिन्यै नमः। ॐ कट्वाङ्गिन्यै नमः। ॐ दीर्घलम्बोदरायै नमः। ॐ मालिन्यै नमः। ॐ त्रियोगिन्यै नमः। ॐ काल्यै नमः। ॐ कङ्कालधारिण्यै नमः। ॐ चक्रिण्यै नमः। ॐ कङ्काल्यै नमः। ॐ भुवनेश्वर्यै नमः। ॐ तालुक्यै नमः। ॐ महामायायै नमः। ॐ यमदूत्यै नमः। ॐ करालिन्यै नमः। ॐ कौशिक्यै नमः। ॐ रोमजङ्घायै नमः। ॐ प्रभातिन्यै नमः। ॐ विशालकर्मणे नमः। ॐ काकदृष्ट्यै नमः। ॐ अधोमुख्यै नमः। ॐ मुण्डाग्रधारिण्यै नमः। ॐ व्याघ्र्यै नमः। ॐ काङ्क्षिण्यै नमः। ॐ प्रेतभूषण्यै नमः। ॐ दुर्जटिन्यै नमः। ॐ विकल्पिन्यै नमः। ॐ कपालिन्यै नमः। ॐ सर्वतोमुख्यै नमः। ॐ चतुष्षष्टिनियोगिनीभ्यो नमः। योगिनीपूजां समर्पयामि। अष्टभैरवपूजां करिष्ये। ॐ असिताङ्गभैरवाय नमः। ॐ क्रोधभैरवाय नमः। ॐ ऋरुभैरवाय नमः। ॐ चण्डभैरवाय नमः। ॐ कपालभैरवाय नमः। ॐ कट्वाङ्गभैरवाय नमः। ॐ उन्मत्तभैरवाय नमः। ॐ भीषणभैरवाय नमः। भैरवपूजां समर्पयामि। अथ अष्टोत्तरशतनामपूजां करिष्ये। ॐ दुर्गायै नमः। ॐ दारिद्र्यशमन्यै नमः। ॐ दुरितघ्न्यै नमः। ॐ दुरासदायै नमः। ॐ लक्ष्म्यै नमः। ॐ लज्जायै नमः। ॐ महाविद्यायै नमः। ॐ श्रद्धायै नमः। ॐ पुष्ट्यै नमः। ॐ सुधायै नमः। ॐ ध्रुवायै नमः। ॐ महारात्र्यै नमः। ॐ महामायायै नमः। ॐ मेधायै नमः। ॐ मात्रे नमः। ॐ सरस्वत्यै नमः। ॐ शिवायै नमः। ॐ शशिधरायै नमः। ॐ शान्तायै नमः। ॐ शाम्भव्यै नमः। ॐ भूतिदायिन्यै नमः। ॐ तामस्यै नमः। ॐ नियतायै नमः। ॐ नार्यै नमः। ॐ काल्यै नमः। ॐ नारायण्यै नमः। ॐ कलायै नमः। ॐ ब्राह्म्यै नमः। ॐ वीणाधरायै नमः। ॐ वाण्यै नमः। ॐ शारदायै नमः। ॐ हंसवाहिन्यै नमः। ॐ त्रिशूलिन्यै नमः। ॐ त्रिनेत्रायै नमः। ॐ ईशानायै नमः। ॐ त्रय्यै नमः। ॐ त्रेतमायायै नमः। ॐ शुभायै नमः। ॐ शङ्किन्यै नमः। ॐ चक्रिण्यै नमः। ॐ घोरायै नमः। ॐ कराल्यै नमः। ॐ मालिन्यै नमः। ॐ मत्यै नमः। ॐ माहेश्वर्यै नमः। ॐ महेश्वासायै नमः। ॐ महिषघ्न्यै नमः। ॐ मधुव्रतायै नमः। ॐ मयूरवाहिन्यै नमः। ॐ नीलायै नमः। ॐ भारत्यै नमः। ॐ भास्वराम्बरायै नमः। ॐ पीताम्बरधरायै नमः। ॐ पीतायै नमः। ॐ कौमार्यै नमः। ॐ पीवरस्तन्यै नमः। ॐ रजन्यै नमः। ॐ राधिन्यै नमः। ॐ रक्तायै नमः। ॐ गदिन्यै नमः। ॐ घण्टिन्यै नमः। ॐ प्रभायै नमः। ॐ शुम्भघ्न्यै नमः। ॐ सुभगायै नमः। ॐ सुब्रुवे नमः। ॐ निशुम्भप्राणहारिण्यै नमः। ॐ कामाक्ष्यै नमः। ॐ कामुकायै नमः। ॐ कन्यायै नमः। ॐ रक्तबीजनिपातिन्यै नमः। ॐ सहस्रवदनायै नमः। ॐ सन्ध्यायै नमः। ॐ साक्षिण्यै नमः। ॐ शाङ्कर्यै नमः। ॐ द्युतये नमः। ॐ भार्गव्यै नमः। ॐ वारुण्यै नमः। ॐ विद्यायै नमः। ॐ धरायै नमः। ॐ धरासुरार्चितायै नमः। ॐ गायत्र्यै नमः। ॐ गायक्यै नमः। ॐ गङ्गायै नमः। ॐ दुर्गायै नमः। ॐ गीतघनस्वनायै नमः। ॐ चन्द्रमयायै नमः। ॐ मक्यै नमः। ॐ छायायै नमः। ॐ चार्वङ्ग्यै नमः। ॐ चन्दनप्रियायै नमः। ॐ जनन्यै नमः। ॐ जाह्नव्यै नमः। ॐ जातायै नमः। ॐ शाम्भव्यै नमः। ॐ हतराक्षस्यै नमः। ॐ वल्लर्यै नमः। ॐ वल्लभायै नमः। ॐ वल्यै नमः। ॐ वल्यलङ्कृतमध्यमायै नमः। ॐ हरीतक्यै नमः। ॐ हयारूढायै नमः। ॐ भूत्यै नमः। ॐ हरिहरप्रियायै नमः। ॐ वज्रहस्तायै नमः। ॐ वरारोहायै नमः। ॐ सर्वसिद्ध्यै नमः। ॐ वरप्रदायै नमः। ॐ श्रीदुर्गादेव्यै नमः। अष्टोत्तरशतनामपूजाः समर्पयामि। सद्गुग्गुल्वगराशिरगन्धादिसुमनोहरं धूपं ग्रहणदेवे च दुर्गे देहि नमोऽस्तु ते। श्रीदुर्गायै नमः। धूपमाघ्रापयामि। पट्टसूत्रलोद्वर्ति गोघृतेन समन्वितं दीपं जानमिदं देवि ग्रहाणप्रियेऽर्पितं। श्रीदुर्गायै नमः। दीपं दर्शयामि। जुषाणदेवि देवेद्यं नानाभक्त्यैः समन्वितं परमान्नं मया दत्तं सर्वाभीष्टं प्रयच्छ मे। श्रीदुर्गायै नमः। नैवेद्यं समर्पयामि। गङ्गादिसलिलोद्भूतं पानीयं पावनं शुभं। स्वादूदकं मया दत्तं गृहाण परमेश्वरी श्रीदुर्गायै नमः। स्वादूदकं समर्पयामि। पूगीफलसमायुक्तं नागबल्यादलीर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिरिक्यतां श्रीदुर्गायै नमः। क्रमुकताम्बूलं समर्पयामि। ॐ जातवेदसे सुनवाम सोममरति यतो निदाहाति वेदाः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले च जुष्टां दुर्गां देवीं चरणमहं प्रपद्ये। सुदरसि दरसे नमः, सुदरसि दरसे नमः। अग्ने त्वं पारयानव्या आत्मां त्वत्तिभिरति दुर्गाणि विश्वा पूश्च वृद्धे बाहुलन अर्वे भवातोकायतनायाय संयोः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननावदूरिताति परशे अग्ने अत्रिवन्नमसा गृणानो अस्माकं वाद्यविता तनूनां प्रतनाजितकं समानमग्रमग्निकं भवेम परमासदत्तात् स नः पर्षदति दुर्गाणि विश्वाच्चमद्देवो अतिदुरितात्यग्निः। मन्त्रे पुष्पाञ्जलिं समर्पयामि। ॐ राजाधिराजाय प्रदक्यदायिने नमः। वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। पर्याप्य अनन्तराय यत्सर्वत्तमतिरात्र उत्तममहर्भवति सर्वस्याप्ते सर्वत्र जित्ते सर्वमेव तेन नोति सर्वं जयति। तं द्रष्टं जनामुभयं समाकृतमत्तभ्यं दत्तामुरोणश्च मन्यो बियन्दधानार्दायेषुत्रावप्राजितासो अपनिलायन्ताम्। ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महीचाः। गोब्राह्मणेभ्यश्चुपमत्तु नित्यं लोकात् समस्ताः सुखिनो भवन्तु। वेदोक्तमङ्गलनीराजनं दर्शयामि। छत्रचामराद्य किल राजोपचारपूजा समर्पयामि। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। प्रसन्नार्घ्यं समर्पयामि। या फलनिरित्यस्य तर्वणो विषघोषदयोऽनुष्टुप कृतस्य कर्मणः साङ्गतफलसिद्ध्यर्थे पूर्णफलहोमे विनियोगः। ಮಾತಿರಲೆ ಪಣ್ಣೆ ಇದಂ ಫಲಂ ಮಯಾ ದೇವ ಹೋಮಿತಂತೆ ಹುತಾಶನ ತೇನ ಮೇ ಸಫಲ ಪ್ರಾಪ್ತಿಃ ಭವೇತ್ ಜನ್ಮನಿ ಜನ್ಮನಿ. ಪೂರ್ಣಾವತಿ ಆಪುಂಡು. पूर्णावतिकालः सुमुहूर्तमस्तु भवन्तो ब्रुवन्तो पूर्णावतिकालः सुमुहूर्तमस्तु। आद्यपात्रमुत्तरतो निधाय परिचि पूर्णपात्रमे दीपानां दृश्यम् ब्रह्माणं मुद्वासयामि। शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु विष्णुमस्तु आयुष्यमस्तु आरोग्यमस्तु शिवं कर्मास्तु कर्मसमृद्धिरस्तु। चण्डिका महाकाली महालक्ष्मी महासरस्वत्यात्मिका चण्डिका दुर्गान्द्रलक्ष्मीरमेश्वर रक्षाप्रसादसिद्धिरस्तु। गोपालनालोप उपदां राजचन्द्राग्निर्देवताग्निप्रस्थाने विनियोगाग्नेय नमः श्रद्धाम्। आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। श्रीगुरुभ्यो नमः। प्रार्थनां समर्पयामि। सिन्दूराभं त्रिनेत्रं पृथुवरजठरं हस्तपद्मीर्ददानं दन्तं पाशाङ्कुशेष्टान्युरुकरविलसद्बीजपूराभिरामं बालेन्दुज्योतिमौलिं करिपतिवदनं दानपूरार्द्रगण्डं भोगीन्द्राबद्धभूषं भजत गणपतिं रक्तवस्त्राङ्गरागं। महागणपतये नमः। प्रार्थनां समर्पयामि। मातर्मे मधुकैटभग्निमहिष प्राणापहारोद्यमे हेलानिर्मितधूम्रलोचनमदे हे चण्डमुण्डार्जिनी निःशेषीकृतरक्तबीजदनुजे नित्ये निशुम्भापहे शुम्भध्वंसनि संहराशु दुरितं दुर्गे नमस्तेऽम्बिके। पूर्णेन्दुप्रतिमद्युतिं निजवतं सेन्दुं शुधाराप्लुतां भक्तानां कृपया कराब्जविलसद्दिव्यायुधैः संयुतां क्रूरारिग्रहभूतभीतिनिवहान् सर्वाशुभान् तत्क्षणात् संहृत्याशु सुदिष्टतामिह महालक्ष्मीं सदा भावये। चण्डिका दुर्गा परमेश्वर्यै नमः। प्रार्थनां समर्पयामि। नमो द्विशीर्ष्णे त्रिपदे चतुःशृङ्गाय तन्तवे सप्तहस्ताय यज्ञाय त्रयी विद्यात्मने नमः। अग्नये नमः। प्रार्थनां समर्पयामि। सर्वक्षेत्रमयो यस्मात् सर्वतीर्थमयो यतः अतो हरिप्रियोऽसि त्वं पूर्णकुम्भ नमोऽस्तु ते। गङ्गा भागीरथ्यै नमः। ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ. ಚಂಡಿಕಾಯಾಗದ ಪೂಜೆದ ಪೂರ್ಣಾಹುತಿದ ಪ್ರಸನ್ನ ಕಾಲೊಡು ನಮ್ಮ ಮಾತ ಒಟ್ಟುಡು ಆ ದೇವಿಡ ಭಕ್ತಿಡು ಶ್ರದ್ಧೆಡು ಪ್ರಾರ್ಥನೆ ಮಲ್ತೊನ್ಗ. ಚಂಡಿಕಾಯಾಗನು ನಮ್ಮ ದೇವರೆಗೆ ಅರ್ಪಣೆ ಮಲ್ಪನಾದ ಪೊರ್ತುಡು ಐಟ್ ಮಸ್ತ್ ಲೋಪದೋಷ ಉಪ್ಪರೆಯಗ್ ಸಾಧ್ಯತೆ ಉಂಡು. ದೇಗ ಪಣ್ಣುಂದಾಂಡ ಕಾಲ ಅಂಚ ಉಂಡು. ನಮಕ್ ಒಂಜಿ ತೆರಿನುಂದಾಂಡ 10 ವಿಷಯ ನಮಕ್ ತೆರಿಯಂದಿನ ಉಂಡು. ಅನೇಡ್ದಾವರ ನಮ ಆ ಮಹಾತಾಯಿಗೆ ಕೊರ್ಪಿನಂಚಿತ್ತಿನ ವಸ್ತು ಒಂಜಿ ಪೂಪರೆಯಾವು ಅಥವಾ ತಾರಾಯಿ ಉಪ್ಪರೆಯಾವು ಪರಂದುಪ್ಪರೆಯಾವು ಐಟ್ ಏತು ದೋಷ ಉಂಡು ಏತು ಲೋಪ ಉಂಡು ಅಂತ ನಮಕ್ ಗೊತ್ತುಜ್ಜಿ. ದೇಗ ಪನ್ನಾಗ ನಮ ಒಂಜಿ ಮನುಷ್ಯಗೆ ಕೊರ್ನಗನೆ ನಮ ಅವೇನು ಏತು ಕ್ಲೀನ್ ಮಲ್ಪೊಡ ಆತ ಕ್ಲೀನ್ ಮಲ್ತದು ದೆಕ್ಕದು ಅಗಲೆಗೆ ನಮ ಕೊರ್ಪ. ಅಂಚಿತ್ತಿನವಲು ದೇವರೇರು ಮಾತ ಶಕ್ತಿನ್ಲ ಮೀರ್ದು ಇಪ್ಪನಂಚಿತ್ತಿನ ಮಹಾತಾಯಿ ಮಹಾತಾಯಿಗೆ ಕೊರ್ಪಿನಂಚಿತ್ತಿನ ವಸ್ತುಡು ನಮ ಏತು ಪರಿಶುದ್ಧ ಮಲ್ತುಂಡಲ ಅವು ಕಮ್ಮಿ ಹಿಂದೆ ನಮಕ್ ತೋಜೋಡು. ಅಂಚಿತ್ತಿನ ಭಾವನೆ ಇತ್ತದು ನಮ್ಮ ಆ ದೇವಿಗೆ ಅರ್ಪಣೆ ಮಲ್ತ ಅಂದಾಂಡ ಅತನಗ ಆ ಮಹಾತಾಯಿ ಅವೇನು ಪೊರ್ಲುಡು ಸ್ವೀಕಾರ ಮಲ್ಪನ ಮುಖಾಂತರವಾದ ನಮಕ್ ಬೋಡಿತ್ತಿನ ಇಷ್ಟಾರ್ಥನ ಕಾಲ ಕಾಲಗು ಪೂರ ಆ ಮಹಾತಾಯಿ ಅನುಗ್ರಹ ಮಲ್ಪೊಲೊಂದು. ದಾಯೇಗ ಬಣ್ಣಗ ಇಡೀ ಪ್ರಪಂಚಗೂ ಅಪ್ಪಿನ ಸ್ಥಾನಡು ಉಪ್ಪುನಾಲ ಅನೆಡ್ದು ಅವರ ಜೋಕುಲೆಗ್ ಒವು ಕಾಲೊಡು ಒವು ವಸ್ತು ಬೋಡ ಅವು ಅಪ್ಪೆ ಅನಾಲೆಗ್ ಖಂಡಿತ ಒಂಜಿ ಗೊತ್ತುಂಡಿ. ಗೊತ್ತುಜ್ಜಿ ಪಣ್ಣಂದಾಂಡ ಅಪ್ಪೆ ಆದುಪ್ಪರಿಗೂ ಸಾಧ್ಯನೇ ಇಜ್ಜಿ ಇಂದರ್ಥ. ಅಪ್ಪೆ ಅಂದಾಂಡ ಜೋಕುಲೆಗ್ ಒವು ವಸ್ತುನು ಕೊರ್ನು ಅಂದಾಂಡ ಎಡ್ಡೆ ಆಪುಂಡು ಒವು ಕಾಲೊಡು ಒವು ಕೊರಡು ಪಣ್ಪಿನಂಚಿತ್ತನ ಖಂಡಿತ ಗೊತ್ತುಂಡು. ಅನೆಡ್ದಾವರ ಆ ಅಪ್ಪೆಡ ನಮ್ಮ ದಾದ ಪ್ರಾರ್ಥನೆ ಮಲ್ಪುನು ಪಣ್ಣಂದಾಂಡ ನಮ್ಮ ಜೀವನೊಡು ಇತ್ತಿನಂಚಿತ್ತಿನ ಕಷ್ಟಲು ದಾದ ಉಂಡು ಅವು ಪೂರ ಪರಿಹಾರ ಆವಡು. ನಮಕ್ ಸುಖ ಮಾತ್ರ ಬೋಡು ಪಂಪಿನಂಚಿತ್ತಿನ ಪ್ರಧಾನ ಉದ್ದೇಶ. ಪ್ರತಿನಿತ್ಯಲ ಎಂಕಲೆಗ್ ಸುಖತೋ ಜೀವನ ಎಂಕಲೆಗ್ ಬೋಡು ಪಂಪಿನಂಚಿತ್ತಿನ ಮಾತೆರೆಗ್ಲ ಒಂಜಿ ಬಯಕೆ. ಆ ಸುಖಕ್ಕೂ ಕಾರಣ ಎಂಚಿತ್ತಿನ ವಸ್ತುಲು ಮಸ್ತ್ ವಿಧವಾದ ಉಪ್ಪರಿಯಾವು. ಅವು ನಮಕ್ ಒಂಜಿ ಇಲ್ಲಡ್ದಾವರ ಸುಖ ಉಪ್ಪರಿಯಾವು ಅಥವಾ ಒಂಜಿ ವಾಹನಡ್ದಾವರ ನಮಕ್ ಸುಖ ಉಪ್ಪರಿಯಾವು ಅಥವಾ ನಮಕ್ ಒಂಜಿ ಜಾಗ ತಿಕ್ಕಿನೇಡ್ದಾವರ ನಮಕ್ ಸುಖ ಉಪ್ಪರಿಯಾವು. ಇಂಚ ಮಸ್ತ್ ವಿಧದ ಸುಖಕ್ಕೂ ಕಾರಣ ಆಯನಂಚಿತ್ತಿನ ವಸ್ತುಲು ಪೂರ ನಮ್ಮ ಜೀವನೋಡು ಒದಗದು ಬರೋಡು. ಅವು ಎಂಚ ಬಣ್ಣಾಗ ಒವು ಕಾಲೊಡು ಒವು ವಸ್ತು ನಮಕ್ ಬರೋಡ ಅಥನಗ ನಮಕ್ ಆ ವಸ್ತು ನಮಕ್ ತಿಕ್ಕೊಡು ಒಂದು. ದಯೇಗ ಬಣ್ಣಗ ಪ್ರಾಯಾಂಡ್ ನನ್ನ ಲಕ್ಕರೆ ಕೂಡುಜಿ ಅಂಚಿತ್ತಿನ ಸಂದರ್ಭೋಡು ನಮಕ್ ಬೈಕ್ ಬತ್ತುಂಡದಾನಿ ಕಾರ್ ಬತ್ತುಂಡದಾನಿ ದಾಲ ಉಪಯೋಗ ಪಂಡ ನಮ್ಮ ಜವನಾದಿಗಡೆ ಉಪ್ಪನಾಗ ನಮಕ್ ನಾಲ್ ದಿಕ್ಕು ತಿರ್ಗರೆಗ್ ಅಥವಾ ನಮ್ಮ ಉದ್ಯೋಗ ಮಲ್ಪರೆಗ್ ಪೋವರೆಗ್ ನಮಕ್ ಬೋಡಿತ್ತಿನ ಆ ವಾಹನ ಪೂರ ನಮಕ್ ತಿಕ್ಕನು ಅಂದಾಂಡ ಅತನಗ ಐಕೊಂಜಿ ಸಾರ್ಥಕ್ಯ ಉಂಡು ಅಂದರ್ಥ. ಅಂಚ ಆ ಅಪ್ಪೆ ನಮಕ್ ಓವು ಕಾಲಡು ಓವು ವಸ್ತು ತಿಕ್ಕನುಂದಾಂಡ ನಮಕ್ ಶ್ರೇಯಸ್ಸಾಪುಂಡ ಅವೇನು ಪೂರ ಆ ಮಹಾತಾಯಿ ಅನುಗ್ರಹ ಮಲ್ಪೊಡು ಪಂಡದು ನಮ್ಮ ಭಕ್ತಿಡು ಪ್ರಾರ್ಥನೆ ಮಲ್ಪುನು. ಈ ಚಂಡಿಕಾ ಯಾಗ ಪನ್ಪಿನಂಚೆತ್ತಿನ ದೇವಿನ ಮಹಿಮೆನು ಕೊಂಡಾಡನಂಚೆತ್ತಿನ ಮಂತ್ರ ಮಾರ್ಕಂಡೇಯ ಪುರಾಣಡು ದೇವಿನ ಮಹಿಮೆನ ಪನ್ಪಿನಂಚೆತ್ತಿನ ಆ ಮಹಾಮಂತ್ರಾರ್ಧಾವರ ನಮ ಇನಿ ಹೋಮ ಮಲ್ತದ. ಆ ದೇವಿನ ಮಹಿಮೆನು ಪಣ್ಣಗ ಒಂಜೊಂಜಿ ರಾಕ್ಷಸರೇನು ಪೂರ ನಮ ಸಂಹಾರ ಮಲ್ಪನಂಚೆತ್ತಿನ ದೇವಿನ ಮಹಿಮೆ ನಮಕ್ ತೂವರೆ ತಿಕ್ಕೊಂಡು ಓಲು ಪಣ್ಣಂದ ಅಂಡ ದೇವಿ ಮಹಾತ್ಮ್ಯ ನಮ ವರ ಆಟ ತೂಯ ಅಂದ ಅಂಡ ದೇವಿನ ಮಹಿಮೆ ಏತಂದು ನಮಕ್ ಗೊತ್ತಾವನು. ಅವೇನೇ ಸಪ್ತಶತಿ ಪನ್ಪಿನಿ ಅಂಚೆತ್ತಿನ ಮಧುಕೈಟ ಬೇರೆನು ಚಂಡಮುಂಡೆರೇನು ಪೂರ ಸಂಹಾರ ಮಲ್ತದು ಲೋಕೋಗು ಇಡೀ ಇಂದ್ರಾದಿ ದೇವತೆಗಳ ಬೋಡೈತ್ತಿನಂಚೆತ್ತಿನ ಸುಖನ ಪೂರ ಆ ಮಹಾತಾಯಿ ಅನುಗ್ರಹ ಮಲ್ತೊಲ್ಗೆ. ಅಂಚನೆ ನಮ್ಮ ಜೀವನೊಡ್ಲ ಒವು ರೀತಿದ ರಾಕ್ಷಸರ್ನಗುಲು ಒವು ರೂಪೊಡು ಬರ್ಪೆರೆಂದು ನಮಕ್ ಗೊತ್ತುಜ್ಜಿ. ನಮ್ಮ ಒಂಜಿ ಇಡೀ ಒಂಜಿ ಭಾರತ ದೇಶ ಅಂದಾಂಡ ಐಕ್ ಏತ್ ರೀತಿದ ಆಕ್ರಮಣ ಆವರೆಗೂ ಸಾಧ್ಯ ಉಂಡು ಒಂದು ನಮಕ್ ಗೊತ್ತುಜ್ಜಿ. ಒವು ವಿಧೊಟ್ಲ ಆವಲಿ ಅಂಚೆತ್ತಿನ ಒವ್ವೇ ಒಂಜಿ ಆಸುರಿ ಶಕ್ತಿ ಇತ್ತನಂದಾಂಡ ಅವೇನು ಪೂರ ಆ ಮಹಾತಾಯಿ ಸಂಹಾರ ಮಲ್ಪಡು ನಮ್ಮ ಇಡೀ ರಾಷ್ಟ್ರಗೂ ಕ್ಷೇಮನ ಕೊರಡು ನಮ್ಮ ಇಡೀ ಪರಿವಾರಗೂ ನಮ್ಮ ಇಡೀ ಭಕ್ತವರ್ಗಗೂ ಮಾತ ಬರ್ಪಿನಂಚಿತ್ತಿನ ಆಪತ್ತೊಲೇನು ದುರಿತೊಲೇನು ಪೂರ ಆ ಮಹಾತಾಯಿ ಪರಿಹಾರ ಮಲ್ಪಡು ಮಾತರೆಗ್ಲ ಬೋಡಿತ್ತನಂಚಿತ್ತಿನ ಇಷ್ಟಾರ್ಥನ ಪೂರ ಆ ದೇವಿ ಅನುಗ್ರಹ ಮಲ್ಪಡು. ಆ ದೇವಿನ ಪೂಜೆ ಮಲ್ತನಂದಾಂಡ ಸ್ತುತಾ ಸಂಪೂಜಿತಾ ಪುಷ್ಪೈ ಗಂಧಧೂಪಾದಿಭಿಸ್ತಥಾ ದದಾತಿ ವಿತ್ತಂ ಪುತ್ರಾಂಶ್ಚ ಮತಿಂ ಧರ್ಮೇ ಗತಿಂ ಶುಭಾಂ ಪಂಡಿಲಕ್ಕನೆ ಆ ದೇವಿನ ಪೂಜೆ ಮಲ್ತಾಂದಾಂಡ ಚಂಡಿಕಾ ಯಾಗ ಮಲ್ತಾಂದಾಂಡ ನಮಕ್ ಬೋಡಿತ್ತಿನಂಚಿತ್ತಿನ ಧನ ಸಂಪತ್ತು ಧಾನ್ಯ ಸಂಪತ್ತನು ವಂಶಾಭಿವೃದ್ಧಿನ ಪೂರ ಆ ಮಹಾತಾಯಿ ಅನುಗ್ರಹ ಮಲ್ಪೋಲ್ಗೆ. ಆತ ಮಾತ್ರ ವಂದೆ ಮತಿಂ ಧರ್ಮಿ ಪಂಡ ಎಡ್ಡೆ ತಾದಿಡು ಪೋವರೆಗೆ ಬೋಡಿತ್ತಿನಂಚಿತ್ತಿನ ಎಡ್ಡೆ ಪ್ರೇರಣೆನು ಆ ಮಹಾತಾಯಿ ಅನುಗ್ರಹ ಮಲ್ಪೋಲು ನಮ್ಮ ಎಡ್ಡೆ ತಾದಿಗೆ ಪೋವರೆಗೆ ಪ್ರೇರಣೆ ಮಲ್ಪೋಲು ಪಂಡದು ಆ ಚಂಡಿಕಾಯಾಗದ ಫಲಶ್ರುತಿ. ಅಂಚ ನಮ್ಮ ಇಡೀ ಗ್ರಾಮದ ಭಕ್ತವರ್ಗ ಮಾತ ಒಟ್ಟು ಸೇರ್ದು ಆ ಮಹಾತಾಯಿನ ಆರಾಧನೆಯನ್ನು ನಮ್ಮ ಮಲ್ತುದ. ಇಂಚನೆ ಮಿತ್ತುಗ್ಲ ಮಾತೆರ್ಗ್ಲ ಬೋಡಿತ್ತಿನಂಚಿತ್ತಿನ ಐಕ್ಯಮತ್ಯನು ಮಾತೆರ್ಲ ಈ ಜಾಗಗೆ ಬತದು ಆ ಮಹಾತಾಯಿನ ಸೇವೆ ಮಲ್ಪರಿಗೆ ಬೋಡಿತ್ತಿನಂಚಿತ್ತಿನ ಸಕಲ ಸಂಪತ್ತನ್ನು ಪೂರ ಆ ತಾಯಿ ಅನುಗ್ರಹ ಮಲ್ಪಡು. ಆತ ಮಾತ್ರ ವಂದೆ ಕ್ಷೇತ್ರದ ಸಾನ್ನಿಧ್ಯ ದಿನೇ ದಿನೇ ಅಭಿವೃದ್ಧಿಯಾವಡು ನನಾತ್ ಭಕ್ತ ಜನರು ಈ ಜಾಗಗೆ ಬರಡು ಜಾಗಗೆ ಬರ್ಪಿನ ಮುಖಾಂತರವಾದ ಅಗಲಗಲ ಇಷ್ಟಾರ್ಥ ಈ ಜಾಗಡು ಸಿದ್ಧಿಯಾಪಿನ ಮುಖಾಂತರವಾದ ಕ್ಷೇತ್ರದ ದಾದ ಒಂಜಿ ದೀಪ ಉಂಡ ಅವು ಪೊರ್ಲುಡು ಉರಿಯಡು. ಆತ ಮಾತ್ರ ವಂದೆ ಮಾತ ಭಕ್ತರೆಗ್ಲ ಬೋಡಿತ್ತಿನಂಚಿತ್ತಿನ ಸುಖ ಸಮೃದ್ಧಿನ ಪೂರ ಆ ಮಹಾತಾಯಿ ಪರಿಪೂರ್ಣವಾದ ಅನುಗ್ರಹ ಮಲ್ತದು ನಡಪೊಡಡು ಪಂಡತು ಚಂಡಿಕಾಯಾಗದ ಪೂರ್ಣಾಹುತಿದ ಪ್ರಸನ್ನ ಕಾಲೊಡು ಮಾತೆರ್ಲ ಭಕ್ತಿಡು ಶ್ರದ್ಧೆಡು ಕೈ ಮುಗಿದು ಪ್ರಾರ್ಥನೆ ಮಲ್ಪಲೆ ಪಣ್ಲೆ ಅಗ್ನಯೇ ನಮಃ. ಶ್ರದ್ಧಾಂ ಮೇಧಾಂ ಯಶಃ ಪ್ರಜ್ಞಾಂ ವಿದ್ಯಾಂ ಬುದ್ಧಿಂ ಶ್ರಿಯಂ ಬಲಂ ಆಯುಷ್ಯಂ ತೇಜಃ ಆರೋಗ್ಯಂ ದೇಹಿ ಮೇ ಹವ್ಯವಾಹನ ದೇಹಿ ಮೇ ಪರಮೇಶ್ವರಿ. ಶ್ರೀಮದ್ರಮಾರಮಣ ಗೋವಿಂದ. ನಮೋ ದೇವ್ಯೈ ಮಹಾದೇವ್ಯೈ ಶಿವಾಯೈ ಸತತಂ ನಮಃ. ನಮಃ ಪ್ರಕೃತ್ಯೈ ಭದ್ರಾಯೈ ನಿಯತಾ ಪ್ರಣತಾಸ್ಮತಾಂ ರೌದ್ರಾಯೈ ನಮೋ ನಿತ್ಯಾಯೈ ಗೌರ್ಯೈ ಧಾತ್ರ್ಯೈ ನಮೋ ನಮಃ. ಕಲ್ಯಾಣ್ಯೇ ಪ್ರಣತಾವೃತ್ಯೈ ಶುದ್ಧೇ ಗೌರ್ಮ್ಯೈ ನಮೋ ನಮಃ. ನೈಋತ್ಯೈ ಭವೃತಾ ಲಕ್ಷ್ಮೀ ಶರ್ವಾಣ್ಯೈ ನಮೋ ನಮಃ. ದುರ್ಗಾಯೈ ದುರ್ಗವಾರಾಯೈ ಸಾರಾಯೈ ಸರ್ವಕಾರುಣ್ಯೈ ಖ್ಯಾತೈ ತಥೈವ ಕೃಷ್ಣಾಯೈ ಧೂಮ್ರಾಯೈ ಸತತಂ ನಮಃ. ಅತಿಸೌಮ್ಯಾತಿರೌದ್ರಾಯೈ ನತಾತ್ತಸ್ಯೈ ನಮೋ ನಮಃ. ನಮೋ ಜಗತ್ಪ್ರತಿಷ್ಠಾಯೈ ನಮೋ ನಮಃ. ಯಾ ದೇವಿ ಸರ್ವಭೂತೇಷು ಮಾತೃರೂಪೇಣ ಸಂಸ್ಥಿತಾ ನಮಸ್ತಸ್ಯೈ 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 ನಮೋ ನಮಃ. ಯಾ ದೇವಿ ಸರ್ವಭೂತೇಷು ಬುದ್ಧಿರೂಪೇಣ ಸಂಸ್ಥಿತಾ. नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सर्वबाधा प्रशमनं त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यमत्तद्वैरविनाशनं सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते दये भद्रायिनो देवी दुर्गे देवी नमोऽस्तु ते। Thank you. ದೇವರೇ ಕಾಣಿಕೆ ಒಂಜಿ ಪಾಡ್ಲ Thank you.